तक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। श्री गुरुभ्यो नमः। सर्वेषाम् अत्र स्वागतम्। अयि भो मान्याः सुरभारती समुपासकाः, अद्य वयं समागताः अस्मिन् सभाङ्गणे। अत्र उपस्थिताः सन्ति विद्वांसः प्रोफेसर रमाकांत पांडे महाभागाः, पुनश्च प्रोफेसर भारत भूषण त्रिपाठी महाभागाः, प्रोफेसर भगवत शरण शुक्ल महाभागाः, प्रोफेसर देवदत्त सरोदे महाभागाः, पुनश्च अस्यां सभायाम् आध्यक्षं वहन्ति प्रोफेसर ललित कुमार त्रिपाठी महाभागाः। आदौ तावत् सर्वेषाम् उपाख्यानं भवति। अस्तु, 20 निमेषपर्यन्तं सर्वेषाम् उपाख्यानं भवति। आदौ प्रोफेसर रमाकांत पांडे महाभागाः स्वस्य विषयं प्रस्तुवन्ति। महोदयस्य विषयः भवति, सम्माननं कुर्मः। अस्तु, आदौ सम्माननकार्यक्रमः प्रचलिष्यते। अस्तु, अहं प्रोफेसर ललित कुमार त्रिपाठी महाभागं कृपया भवन्तः प्रोफेसर भगवत शरण शुक्ल महोदयं सम्मानयन्तु। अस्तु, श्री महोदय। प्रोफेसर रमाकांत पांडे महाभागाः। प्रोफेसर भारत भूषण त्रिपाठी महाभागाः। करताडनेन सर्वेषाम् अभिनन्दनम्। अस्तु, शाल् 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 शाल्। सर देवदत्त सरोदे महाभाग। सर्वै निवेदनमस्ति, पुनः करताडनेन सर्वेषां स्वागतं भवतु। इदानीं वयं साक्षात् उपाख्याने प्रविशामः। आदौ प्रोफेसर रमाकांत पांडे महाभागाः महोदयस्य विषयः भवति शब्दशास्त्रीय कतिपय सिद्धान्तानां विमर्शः इति। अहं निवेदयामि, कृपया 20 निमेषं यावत् एतस्य विषये कृपया भवन्तः आख्यानं दास्यन्तु। व्याख्यानम्। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यः, नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। जयत्यति बलो रामो लक्ष्मणश्च महाबलः, राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कौशलेन्द्रस्य रामस्याक्लिष्टकर्मणः, हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं, बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। परम श्रद्धेयाः मान्यमान्याः
संस्थानस्यास्य निदेशकाः अस्माकम् अग्रजाः अस्याः विद्वत्संगोष्ठ्याः अध्यक्षाश्च पंडितप्रवराः आचार्याः ललितकुमार त्रिपाठीवर्याः काशीतः समागताः अस्माकम् अग्रजाः परम श्रद्धेयाः विद्वत्तल्लजाः व्याकरणशास्त्रे प्रख्यात यशसः आचार्याः पंडिताः भगवत् शरण शुक्ल श्री महाभागाः अस्मिन्नेव क्रमे अधिमंचम विराजमानाः अस्माकम् अनुजाः अत्यन्तं प्रेष्ठाः विनम्राश्च परमोदाराः व्याकरणशास्त्रे कृतभूरि परिश्रमाः आचार्याः भारतभूषण त्रिपाठीवर्याः एवमेव क्रमे अधिमंचम विराजमानाः देवदत्त सरोदे महाभागाः प्रख्यात यशसः स्वशास्त्रे कृतभूरि परिश्रमाः मम सम्मुखे उपस्थिताः कोणेभ्यः देशस्य समागताः विद्वत्तल्लजाः पंडिताः भगिन्यः मातरः विशेषतः संस्थानस्यास्य गरिष्ठाः छात्राः काशीतः समागताः छात्राश्च संपृक्तेव काशीतः अहम् आगतोऽस्मि। मार्गे मया पृष्टं मदीयं व्याख्यानं कदा तदा आशीष महोदयेन उत्तरितम् 11 वादनतः भवतां व्याख्यानं किन्तु महत् सौभाग्यं प्रागेव अस्माभिः कालः व्याख्यानाय प्राप्तः इति भगवतः विश्वनाथस्य महती कृपा मयि वर्तते। भगवतः विश्वनाथस्य किमप्यपूर्वं प्रसादं गृहीत्वा अहमत्र समागतोऽस्मि। अनुदिनं व्याकरणशास्त्रं वयं पठामः पाठयामश्च। व्याख्यानस्य कृते विषयः मया संस्थानेभ्यः प्रदत्तः। शब्दशास्त्रे कतिपय सिद्धान्तानां विमर्शः इति विषयः मया सद्यः एव दत्तः। भवन्तः जानन्ति व्याकरणशास्त्रं गभीरं शास्त्रम् अत्यन्तं विशिष्टतमं च। अन्य शास्त्रापेक्षया व्याकरणशास्त्रं वैशिष्ट्यं बिभर्ति। यः खलु व्याकरणं सम्यक्तया जानाति अवश्यं सर्वेषु शास्त्रेषु तेषां प्रभावः। यदि अन्यत् किमपि शास्त्रं जानाति किन्तु व्याकरणशास्त्रं सम्यक्तया नैव अवगच्छति मन्येऽहं तस्य प्रभावः व्याकरणं विना तत् शास्त्रेषु तस्य प्रभावः न तादृशः दरीदृश्यते। अतः अवश्यं सर्वैः व्याकरणम् अध्येयम्। व्याकरणशास्त्रे खलु विशिष्टाः सिद्धान्ताः सन्ति। तेषां सिद्धान्तानां संकलनं कथं मनसि आगतम्। काश्यां जुलाई मासे समग्रापि लघु सिद्धांत कौमुदी नत्वा सरस्वतीम् इत्यतः आरभ्य शास्त्रान्तरे प्रविष्टानाम् इत्यन्तं समग्रा लघु सिद्धांत कौमुदी मया अध्यापिता। समग्रापि प्रौढ़ मनोरमा अजंत पुल्लिंग प्रकरणतः अव्ययीभाव समासं यावत् अध्यापनं मया विहितं तत्र कक्षायाम्। अनेके सिद्धान्ताः तत्तत् अध्यापने समागताः। तत्सर्वं समालोच्यैव मन्मनसि एवं भूतः विषयः आगतः।
यं विषयम् आश्रित्य व्याख्यानं कर्तुम् अहमत्र उपक्रमे। यदा प्रौढ़ मनोरमायां गच्छामः बहुविधानि सूत्राणि, तेषु सूत्रेषु नैके सिद्धान्ताः यदा प्रौढ़ मनोरमायां गच्छामः सद्यः एव सूत्रम् आगच्छति हलन्त्यमिति। तत् सूत्रे दीक्षितस्तावत् प्रतिजानीते, प्रतिज्ञां करोति। कथं त्रयः कल्पाः तैः समुद्भाविताः। किमर्थं त्रयः कल्पाः तैः समुद्भाविताः? अन्योन्याश्रय दोष परिहर्तुं, सम्प्रति सिद्धान्तम् उपस्थापयितुं त्रयः पक्षाः तैः गृहीताः। सः कथयति तन्त्रावृत्ति एकशेषान्यतममस्तु इति सिद्धान्तवाक्यम्। एतद् वाक्य विस्फोरणमन्तरा व्याकरणे प्रवेशो न भविष्यति। सः कथयति यदि तंत्रेण कार्यं प्रचलेत किमर्थं लघीयसी आवृत्तिः कर्तव्या भवति। यदि एकशेषेण कार्यं प्रचलेत तदा किमर्थं तावत् संपूर्ण सूत्रस्य आवृत्तिः क्रियते। यदि आवृत्तिः आवश्यकी एव तदा अन्त्य शब्देन कथं भूतः अपराधः आचरितः यस्य तस्य आवृत्तिः क्रियते। दोषस्तु हल पदार्थे तस्य ज्ञानं नास्ति, तत्पदार्थकं बोधकं यत् शब्द स्वरूपं तस्य आवृत्तिः क्रियताम्, अन्त्यस्य आवृत्तिः कथं क्रियते, तेन किम अपराध्यम्। यदि तद्दोष परिहर्तुम् एक देशस्य आवृत्तिः तदा हल इत्यस्य आवृत्तिः क्रियताम्, तदा मध्ये खलु तिष्ठन् कश्चित् जिज्ञासुः पृच्छति यदि एक देशस्य आवृत्तिः क्रियते तर्हि विभक्तेः निर्देशः अवश्यं कर्तव्यः। तत्र का विभक्तिः तत्र भविष्यति। यदि समग्रं सूत्रं भवति तदा समासेन भाव्यं भवति। तत्र समासः खलु दृश्यते। हलियन्त्यमिति एकः पक्षः, हलहान्त्यमिति अपरः पक्षः, औचित्यानौचित्य विचारः क्रियते। किन्तु यदि एकदेशस्य आवृत्तिः क्रियते, हल इत्येव क्रियते, तदा तदुत्तर का विभक्तिः भविष्यति। यदि प्रथमा विभक्तिः हलिति प्रथमान्तं तदा अन्तेन साकं यदि अनुवृत्तिः अन्त्यस्य आगच्छति तदा तेन साकं कथं समन्वयः। यदि अनुवृत्तिः न आगच्छति तर्हि प्रथमान्तस्य आवृत्तिभूतस्य हलित्यस्य पदस्य कोऽर्थः इति दीक्षितस्य समक्षं महती समस्या विद्यते। दीक्षितस्तावत् तां समस्याम् अंगीकृत्य इदानीं सूत्रार्थं करोति। सः कथयति हस्यला इति सूत्रस्य अर्थः क्रियताम्। हस्यला इति सूत्रस्य अर्थः क्रियताम्। यदि हस्यला इति सूत्रार्थः क्रियते तत्रापि प्रश्नः, हकारोत्तरा षष्ठी दृश्यते, तस्याः षष्ठ्याः कः अर्थः। यदि षष्ठी शेषे सूत्रं प्रवर्तते तदा कारक प्रातिपदिकार्थ व्यतिरिक्तः शेषः। यदि कारक प्रातिपदिकार्थ व्यतिरिक्तः शेषः संबंधः तर्हि अत्र संबंधः कः। यदि संबंधः नास्ति, कश्चन विशेष संबंधः नैव निश्चीयते, तदा अपरा समस्या आगमिष्यति। षष्ठी स्थाने योगा सूत्रस्य प्रवृत्ति रूपा समस्या। एतस्य सूत्रस्य प्रवृत्ति अवसरः समागतः। कथमिति किम अनिर्धारितं संबंधमाश्रित्य परिभाषा सूत्रं तत् प्रवर्तते इति। यदि अनिर्धारितं संबंधम् आश्रित्य प्रवर्तते तदा तत्सूत्र वृत्तौ अनिर्धारित पदं नास्ति। नहीं पाणिनिना अनिर्धारिता षष्ठी स्थाने योगा इति सूत्रं विरचि, तदा कथं ज्ञायते अनिर्धारित संबंध विशेषाया षष्ठी सा षष्ठी स्थाने नैव योगा बोध्या इति कथं ज्ञायते। तत्र अनिर्धारित बोधकं पदं नास्ति।
तर्हि तत्सर्वं विचार्यं किमर्थम् इयं परिभाषा इति। संबंध विशेषस्य निर्धारणं केन भवति? मया उक्तं भवतां समक्षं राज्ञः इति। भवद्भिः केनचित् उक्तं राज्ञः इत्यत्र षष्ठी जन्यजनक भावः कथं निश्चीयते? न हि निश्चायकः कश्चन पदार्थः जेन पदार्थेन राजपदोत्तर षष्ठ्याः अर्थ निर्धारणं स्यात्। यदि जन्यजनक भावः उच्यते तदा स्वस्वामी भावोऽपि प्राप्तः। कश्चनपि सम्बन्धः विशेषः तत्र निश्चितः नास्ति। सर्वेपि सम्बन्धाः प्राप्ताः। राज्ञः इत्युक्ते नैके सम्बन्धाः प्राप्ताः। जन्यजनक भावः, स्वस्वामी भावः, आधाराधे बहवः सम्बन्धाः क्रमशः प्राप्ताः। प्राप्तेषु नैकेषु सम्बन्धेषु कः सम्बन्धः स्यात् इति निर्धारयितुं तत्र अनियोगी बोधकं किमपि पदं तत्पदेन उपस्थापितः कश्चन पदार्थः आवश्यकः। यदि अनियोगी बोधकं पदमस्ति तत्पदेन उपस्थापितः पदार्थः तत्र प्रतीयते तदा तत्पदार्थद्वारैव तत्पदोत्तर षष्ठ्याः अर्थ निर्धारणं कर्तुं शक्यम्। यदि पुत्रः इति अनियोगी पदं, राज्ञः इति पदोत्तरं पुत्रः इति पदं, तदा पुत्र पदार्थं विलोक्य राजपदोत्तर षष्ठ्याः अर्थ निर्धारणं कर्तुं शक्यम्। अत्र जन्यजनक भावः। किं वा पुरुषः इति अनुयोगी बोधकं पदं, तदा तत्पदेन उपस्थापितं पदार्थं विलोक्यैव राजपदोत्तर षष्ठ्याः अर्थ निर्धारणं कर्तुं शक्यते स्वस्वामी भावः। तर्हि अनेन व्याख्यानेन व्याकरणे इदं सिद्धं भवति यत् कश्चन अनियोगी बोधक पदजन्य उपस्थापितेनैव पदार्थेन प्रतियोगी पदोत्तर जायमानायाः षष्ठ्याः अर्थ निर्धारणं भवति इति व्याकरणेन अयं सिद्धान्तः आगतः। अयं सिद्धान्तः कतिपय सिद्धान्तेषु अयं सिद्धान्तः आगतः। यदि अनियोगी बोधक पदजन्य पदार्थोपस्थिति द्वारा प्रतियोगी बोधक पदोत्तर जायमानायाः षष्ठ्यार्थ निर्धारणम् इति चेत् तदा इको एणचित्यस्मिन् सूत्रे एक पदोत्तर षष्ठी वर्तते, तत्र अनियोगी बोधकं पदं न दृश्यते। किंतु कश्चन जिज्ञासुः मध्ये आगतः ब्रवीति यणिति अनियोगी बोधकं पदं तत्पदोपस्थापित पदार्थद्वारैव अर्थ निर्धारणं क्रियताम्। केनचित् विदुषा बहुभिः व्याख्याकृतिभिश्च तट्टीकासु अनियोगी बोधक पदेन यण पदं गृहीत्वा विचारः तैः क्रियते, किंतु मद्दृष्ट्या तत् समीचीनं नास्ति। कथमिति तत्प्रसंगमपि अहम् उपस्थापयिष्यामि। कैः टीकाकृतिभिः एवं भूतम् व्याख्यानं कृतं कुत्र कुत्र टीकासु, तदपि अहम् अत्र उपस्थापयिष्यामि। प्रथमं तावत् तस्य उपरि विचारः क्रियते यः उत्पत्स्यमानः पदार्थः, यः खलु पदार्थः उत्पत्स्यमानः, सः उत्पत्स्यमानः यः पदार्थः सः पदार्थः न हि प्रतियोगी वाचक पदोत्तर षष्ठ्याः अर्थ निर्धारणं कर्तुं शक्नोति। कथम इदानीं सः अस्तेव नहि स तु उत्पत्स्यमानः। यण पदार्थस्तु उत्पत्स्यमानः विद्यते। यदि उत्पत्स्यमानं पदार्थं स्वीकृत्य षष्ठ्याः अर्थ निर्धारणं क्रियते तदा एते सर्वेपि छात्राः इदानीं पितरः सन्ति एवं भूतः व्यवहारः भविष्यति। एते कथयिष्यन्ति नाहं पिता इति, मम पार्श्वे इदानीं विवाहः अपि नास्ति, पुत्रः नास्ति, कथमहं पिता? तदा अहं कथयिष्यामि अग्रे विवाहो भविष्यति, एवं च पुत्रः उत्पत्स्यमानः, तादृशम् उत्पत्स्यमानं पुत्रमाश्रित्य सम्प्रति भवान् पिता इति व्यवहारः क्रियते। किन्तु एतावान् व्यवहारः लोके न दरीदृश्यते। उत्पत्स्यमानं पदार्थम् आश्रित्य न भवति तत्र षष्ठ्याः निर्धारणम्। अतः यण इति उत्पत्स्यमानः। इदानीं यण उत्पत्स्यमानो विद्यते, अतएव विधेयः। यदि अयम् उत्पन्नः स्यात् पूर्वतः एव सिद्धः स्यात् तदा अयं विधेयः न स्यात्।
यतः अयं विधेयः अपूर्वः अतएव उत्पत्समानः भविष्यमाणः भविष्यमाणं पदार्थम् उररीकृत्य प्रतियोगिवाचक पदोत्तर षष्ठ्याः अर्थ निर्धारणं कर्तुं सर्वथा दुस्सकम्। एतावता इदानीं एक पदोत्तर षष्ठ्याः अर्थः यः सम्बन्धः सामान्यः तत्र विशेष संबंधः इदानीम् अनिर्धारितः। यदि विशेषः संबंधः अनिर्धारितः तदा इदं निश्च प्रचम जातम् यत् षष्ठी स्थाने योगासूत्रस्यास्य प्रवृत्ति बीजम् अनिर्धारित संबंध विशेषभूतम् इति अयं सिद्धान्तः सम्प्रति आगतः। तादृशमेव सिद्धान्तं दीक्षितेन मनसि कृत्य उक्तं वृत्तौ अनिर्धारित संबंध विशेषाया षष्ठी सा स्थाने नैव योगाबोध्या इति एतादृशं सिद्धान्तं स्वीकृत्य दीक्षितेन तत्र उक्ता रीतिः। किंच यदि स्थाने आगच्छति इकः स्थाने इति भवति तदा वक्तव्यम् स्थान पद समभिव्यहारेण कथं ज्ञायते यत्र संबंधः विशेषः अयं संबंधः अत्र संबंध विशेषस्य प्रतीतिः कथं भविष्यति। आगच्छतु स्थानपदम् तदा दीक्षितस्तावत् प्रतिजानीते अत्रापि स्थानं प्रसंगः। सिद्धांत कौमुदी अत्यंतं सरल भावनया अहं ब्रवीमि। एकमेव सिद्धांतं सम्प्रति अग्रे गच्छामि। बहवः सिद्धान्ताः सन्ति तर्हि सः कथयति स्थानमिति प्रसंगः। स्थानमिति प्रसंगः तर्हि स्थानपदजन्या उपस्थितिः प्रसंगपदार्थस्य तत्पदार्थेन किम् एक पदोत्तर षष्ठ्याः निर्धारणं भविष्यति। तदा टीकाकृद्भिः उच्यते प्रसंगः इति प्राप्तिः। किं प्राप्ति पदार्थेन तन्निर्धारणं कर्तुं शक्यते तदा प्राप्तिः अत्र ज्ञानमिति। अतएव एक विषयके ज्ञाने यदि एक विषयकं ज्ञानम् अजाव्यवहित पूर्वत्व विशिष्टं चेत् तदा ज्ञान उत्पन्नो भविष्यति। तः अजाव्यवहित पूर्वत्व विशिष्टम एक विषयकं ज्ञानम जत् तत् ज्ञानम भ्रमः। यदि अजाव्यवहित पूर्वत्व विशिष्ट एक विषयकं ज्ञानम प्रमात्मकं स्यात् प्रयोक्तव्यं स्यात् तदा सर्वेपि जनाः लोके व्यवहारं करिष्यन्ति। किं सुधी उपास्यः इति प्रयोगं करिष्यन्ति। सुधी उपास्यः इत्याकारकं यत् शब्द समुदाय स्वरूपं समस्तं पदं विद्यते तत्र अजाव्यवहित पूर्वत्व विशिष्टम एक विषयकं ज्ञानं तत्र विद्यते किंतु तद् ज्ञानं प्रयोक्तव्यं नास्ति व्यवह्रियमाणमपि तद् ज्ञानं नास्ति। अतः सूत्रम् अग्रे गच्छति। सः कथयति यदि एतादृशम् एतद् विषयकं ज्ञानं तदा तत्र ज्ञान विषयकं ज्ञानं कार्यम्। यदि ज्ञान विषयकं ज्ञानं विना एतादृशस्य ज्ञानस्य व्यवहारः लोके क्रियते तदा लोक व्यवहारः सर्वथा असाधुः भविष्यति। अतः तत्र यण विषयकं ज्ञानं कार्यम्। यदि यण विषयकं ज्ञानं तत्र क्रियते तदैव सूत्रं तावन् निर्दिशति अस्मान् प्रयोक्तव्यम्। तदा शुद्ध्युपास्यः इत्यस्य प्रयोगः क्रियते। अतः सूत्र द्वारा बहूनि ज्ञानानि अस्माभिः प्राप्यन्ते। यत् प्राथमिकं ज्ञानं तच्च ज्ञानं सर्वथा परमात्मकं नास्ति। द्वितीयं यद् ज्ञानं तज् ज्ञानं सर्वथा परमात्मकं। तृतीयं यद् ज्ञानं भवति तदा प्रयोक्तव्य रूपं ज्ञानं भवति तस्य प्रयोग अस्माभिः क्रियते। तर्हि व्याकरणस्य एवं भूतः सिद्धान्तः। यदि एवं भूतः सिद्धान्तः निश्चितः जातः तदा हस्सला इत्यत्र हकार पदोत्तर षष्ठ्यर्थः कः भविष्यति। नहीं तत्र कश्चन अनियोगी यह सोपस्थित पदार्थ द्वारा षष्ठ्यर्थं निर्धारयेत। अतः षष्ठी स्थाने योगा सूत्रस्य प्रवृत्ति अवसरः आगतः। यदि प्रवृत्ति अवसरः आगतः
तदा दीक्षितस्तावत् सशंकितो भवति। मनोरमायां सशंकितः दीक्षितः सद्यः एव वदति। किं वदति? सामीप्यं षष्ठ्यर्थः। अयं सिद्धान्तः कतिपय सिद्धान्त विमर्शः। एतस्मिन् सिद्धान्ते विमर्शः कार्यः। अच्छा, दीक्षितस्तावद् ब्रूते किं सामीप्यं षष्ठ्यर्थः। तदुपरि दीक्षितेन कुत्रापि किमपि नोक्तं, केवलं प्रतिज्ञातं सामीप्यं षष्ठ्यर्थः। यदि सामीप्यं षष्ठ्यर्थः तदा यदि नागेशः न स्यात् तदा सामीप्य षष्ठ्यर्थः इति सिद्धान्तः सर्वत्र स्यात्। नागेशस्तावत् सामीप्यं षष्ठ्यर्थः इति प्रतीकं गृहीत्वा न हि दीक्षितम् अनुवदति, तद् भिन्नमेव व्याख्यानं करोति। सः कथयति हस्सलः इति व्याख्याने गुणानां च परार्थत्वात् इति न्यायेन षष्ठी स्थाने योगा इत्यस्य प्रवृत्तिः इति नागेशस्य वाक्यम्। यद्यपि दीक्षितः कथयति सामीप्यं षष्ठ्यर्थः, सम्बन्धः निर्धारितः, परिभाषायाः प्रवृत्ति अवसरः नास्ति, किन्तु नागेशः तम अश्रुत्वैव तम अज्ञात्वैव सः कथयति षष्ठी स्थाने योगा इत्यस्य प्रवृत्तिः कथं गुणानां च परार्थत्वात् इति न्यायेन। गुणानां च परार्थत्वात् एतस्मिन् न्याये तत्र पंचम्यन्त पदद्वयम्, परार्थत्वात् इति एकं पदं, समत्वात् इति द्वितीयं पदं। तर्हि परार्थत्वादि इति हेतुना कस्य सिद्धिः क्रियते, समत्वाद् वा इति हेतुना कस्य सिद्धिः क्रियते। तर्हि परार्थत्वादि इति हेतुना गुणत्वस्य सिद्धिः क्रियते। संज्ञा सूत्राणि परिभाषा सूत्राणि गुणीभूतानि कथं परार्थत्वात् विद्युपकारकत्वात्। यतः गुणीभूतत्वम् एतेषाम् अतएव समत्वम्, यतः समत्वम् अतः संबंधाभावः, अनयोः संबन्धः न भवति। एतद्दिशा नागेशः हस्तला इत्यत्र षष्ठी स्थाने योगा इति सूत्रस्य अप्रवृत्तिं करोति। किन्तु नागेशेन एकं शीर्षकं तत्र दत्तं, सामीप्यं षष्ठ्यर्थः संभवति न वा। तत्र ये भवतां मुख्याः सिद्धान्ताः प्रथमं तान् उपस्थापयन्ति चेत् सर्वे उपकृताः भवन्ति। अतः प्रथमं सिद्धान्तान् वदतु, अनन्तरम् आनुषङ्गिकान् विषये, यतोहि समयः अग्रिमं सत्रमपि वर्तते। जी जी। तर्हि एवं रीत्या अमुं सिद्धान्तम् अत्रैव विभिच्य समाप्य च अग्रे केवलं स्थालीपुलाकन्यायेन अहं तत्र गच्छामि। भवद्भिः कदाचित् श्रुतं व्याकरणशास्त्रे अपरम् एकं नूतनं तथ्यम् उपस्थापयामि। तत् तथ्यं सर्वथा मृग्यं सर्वैः। तच्च तथ्यं किमिति भवद्भिः श्रुतं कर्मणि द्वितीया इति सूत्रे। तत्सूत्रस्य वृत्तौ सर्वैरेव उच्यते वैयाकरणैः अनुक्ते कर्मणि द्वितीया स्यात् इति। अनुक्ते इति यद् विशेषणम् आगतं तस्य विशेषणस्य सार्थक्यं वैयर्थ्यं वा एतस्मिन् सन्दर्भे विशिष्टं सिद्धान्तमहम् उपस्थापयिष्यामि। नागेशस्तावत् तत्र ब्रूते। नागेशः कथयति कर्म द्विविधं भवति, एकम् उद्भूत शक्तिमत् कर्म, अपरञ्च अनुद्भूत शक्तिमत् कर्म इति। कर्म द्विविधं भवति। आचार्येण पाणिनिना एकमेव सूत्रं द्वितीया विधायकं कर्मणीति द्वितीया। तत्तच्छूत्रेषु नैकेषु सूत्रेषु विधीयमानं कर्म एकविधं। कर्तुरीप्सितमं कर्म सूत्रेण कथितं च तथा युक्तं च अधिसिंह गतिबुद्धि। येन केनापि सूत्रेण विधीयमानं कर्म एकविधं। यदि कर्म भिन्नं भिन्नं स्यात् तदा तत्तत् द्वितीया विधायकं सूत्रमपि भिन्नं भिन्नं स्यात्। तो सूत्रस्य वैविध्यं न दरीदृश्यते। एतावता निश्चितं जातं यत् तत्तत् सूत्र प्रतिपादितं यत् कर्म तत्सर्वम् एकविधम्। किन्तु नागेशः कथयति कर्मणि द्वितीया इति सूत्रे कर्म द्विविधम्। एकम् उद्भूत शक्तिमत्,
एकम अनुद्भूत शक्तिमत। कथं ज्ञायते? अत्रत्यं कर्म उद्भूत शक्तिमत, अत्रत्यंच कर्म अनुद्भूत शक्तिमत। देवदत्तः कटं करोतीति कटमित्यत्र उद्भूत शक्तिमत कर्म क्रियते कटः अनेन इत्यादौ कट पदेन यस्य कर्मणः प्रतीतिः तच्च कर्म अनुद्भूत शक्तिमत कर्म इति कथं सर्वं ज्ञायते। तदर्थम एकं सिद्धांतं नागेशः उपस्थापयति। यस्य सिद्धान्तस्य मम शीर्षके प्रवेशः, तत्र बहवः विचाराः सन्ति, किन्तु संक्षेपेण अहं ब्रवीमि। तच्च सिद्धान्तभूतं तत्त्वं नागेशः कथयति शब्द शक्ति स्वभावात् एकम एव हेतुं नागेशः उपस्थापयति। कटं करोति इति वाक्ये कटपदेन उद्भूत शक्तिमत् कर्म प्रतिपाद्यते। कटः क्रियते इति वाक्ये कटपदेन अनुद्भूत शक्तिमत् कर्म प्रतिपाद्यते। किं कारणं? तदेव कटं। कटं तु कट इत्याकारकं प्रातिपदिकं तदेव। यदि तदेव प्रातिपदिकं तर्हि तत्पदेन प्रतिपादितं कर्म भिन्नं भिन्नं कथं भवति? वैविध्ये को हेतुः? तदा नागेशस्य पार्श्वे नास्ति किमपि अन्यदुत्तरमासीत्। मूलकृता किमपि नोक्तं, मौनम् अवलम्बते मूलकारः। किन्तु नागेशः वदति शब्द शक्ति स्वभावात्। विचारयन्तु, शब्देपि काचित् शक्तिः, तस्याः शक्तेः अपूर्व प्रभावः स्वभावः। यथा मनुष्याणां स्वभावः भवति, अस्माकं स्वभावः, भवतां स्वभावः। केषाञ्चित् स्वभावः लेखने, केषाञ्चित् स्वभावः पठने, केषाञ्चित् स्वभावः मनने, केषाञ्चित् स्वभावः श्रवणे। यथा मनुष्याणां स्वभावः भिन्नः भिन्नः भवति, तादृशः तदवत् शब्दानामपि स्वभावः भिन्नः भिन्नः। किन्तु सामर्थ्यस्य स्वभावः, शब्दगताया शक्तिः, शब्दस्य यत् सामर्थ्यं तस्य सामर्थ्यस्य अयं स्वभावः। तत्स्वभावेन अत्र कटं करोति इत्यादौ कटपदेन उद्भूत शक्तिमत् कर्म प्रतिपाद्यते। यदि उद्भूत शक्तौ शक्तिमत् यत् कर्म तस्मिन् कर्मणि द्वितीया भवति शब्द शक्ति स्वभावात्, तदा अनभिहिताधिकारे इति सूत्रं किं करिष्यति? कोपयोगाय तस्य अधिकारस्य, अनभिहिताधिकारस्य। तदा नागेशः इदानीम् एकमेव संक्षिप्तम् उत्तरं ददाति। सः कथयति केवलम् एतस्मिन् सन्दर्भे अभिधान विषये अनभिहिताधिकार सूत्रं तात्पर्यग्राहकम्। एवं रीत्या भवन्तः सर्वे विद्वांसः सन्ति, नाहम् अधिकं वच्मि, अत्यन्तं दूरतः समागतोऽस्मि। तर्हि संक्षिप्तं सिद्धान्तम् अहम् उपस्थापितवान्। कर्म विषयकं सिद्धान्तम् उपस्थाप्य अग्रे मम शीर्षके कश्चन अन्यः खलु सिद्धान्तः आगतः व्याकरणस्य। भवद्भिः दृश्यते, भवन्तः कथयन्ति वयं लक्षणैकचक्षुष्काः, भवन्तः एव कथयन्ति। आचार्याः ये सन्ति ते लक्षैकचक्षुष्काः, वयं लक्षणैकचक्षुष्काः। लक्षणमेव अस्माकं चक्षुः। ये ऋषयः सन्ति, तपस्विनः सन्ति, तेषां चक्षुः लक्ष्यमेव। ये असमत्सदृशाः जीवाः सन्ति, तेषां चक्षुः केवलं लक्षणं। लक्षणं यत् कथयति
तदनुसारम अस्माभिः कार्यं क्रियते। भवतां पार्श्वे पदद्वयम्, अहमत्र पदद्वयं प्रक्षिपामि। एकं पदं रामेण, द्वितीयं पदम् आदर्शेन। उभयत्रापि विभक्तिः, तृतीयान्तं पदम् उभयत्रापि। रामेण इत्यत्र नकारस्य स्थाने अणकारो दृश्यते, किंतु आदर्शेन इत्यत्र नकारो दृश्यते। अत्र कः सिद्धान्तः? अयं सिद्धान्तः कुतः आगतः? यदि उच्यते रामेण इत्यत्र नकारस्य स्थाने अणत्व विधायकं सूत्रम् अट्कुप्वांग नुम व्यवायेपि, तर्हि आदर्शेन इत्यत्रापि अट्क वर्ग पवर्ग आंग नुम एतत् सर्वेषां वर्णानां व्यवधानम् अत्रापि वर्तते। यथा अधिकं प्रविष्टं न तद्धानिः। यदि भवतां पार्श्वे रूपकद्वयम् आवश्यकं, चत्वारि रूपकाणि भवेयुः न तद्धानिः। तथैव यदि अणादिकर्तृक व्यवधान विशिष्टातिरिक्त व्यवधानम् अस्ति तदा अस्तु नाम का क्षतिः। तर्हि कथं ज्ञायते सूत्रेण अयं सिद्धान्तः कथम् आगच्छति यत् आदर्शेन इत्यत्र नकारः दृश्यते, रामेण इत्यत्र अणकारो दृश्यते। अयं सिद्धान्तः कुतः समागतः? तदा तस्य सिद्धान्तस्य विस्फोरणाय ग्रन्थाः अध्येतव्याः। सर्वे ग्रन्थं पठन्ति, किन्तु शास्त्र वासना भिन्ना भिन्ना। यस्य पुरुषस्य यादृशी शास्त्र भावना तस्य पुरुषस्य तादृशः सिद्धान्तः। तो शास्त्र वासना अनुसारमेव व्युत्पत्तिं करोति आचार्यः। तर्हि अट्कुप्वांग नुम विवाहेपि सूत्र व्याख्या अवसरे व्याकरण शास्त्री वासना वासिताः येषाम् अंतःकरणाः तथा भूताः आचार्याः भगवन्तः पतञ्जलयः महाभाष्यकाराः ते कथयन्ति अट्कुप्वांग नुम व्यवायेपि। अत्र पदद्वयम्, अट्कुप्वांग नुम व्यवाये इति एकं पदम्, अपि इति अपरं पदम्। समग्रं सूत्रम् अनुवर्तते। एतस्मात् सूत्रात् यत् पूर्वं सूत्रं किं रसाभ्यां नोण समानपदे, तर्हि रसाभ्यामपि आगच्छति, नकारोपि आगच्छति, अणकारोपि आगच्छति, समानपदेपि आगच्छति। तर्हि एकं रसाभ्यां नोण समानपदे, अपरम अट्कुप्वांग नुम विवाहेपि इत्याकारकं पदं वाक्यम्। अनयोः वाक्ययोः कथं संसर्गः? किंच वाक्य घटकानां पदानां तत्पदेन उपस्थापितानां पदार्थानां कथं विशेष विशेषण भावः इति विचार प्रसंगे तत्र सर्वप्रथमम् अट्कुप्वांग नुम विवाहेपि सूत्रस्य पद विच्छेदो कार्यः। पद विच्छेदः कार्यः कथमिति टीकाकारैः उच्यते। अट च कुश्च पुश्च आंग च नुम च इति अट्कुप्वांग नुमः इति टीकाकृतभिरुच्यते। अट च कुश्च पुश्च आंग च नुम च इति अट्कुप्वांग नुमः। ऐर्व्यवायः अट्कुप्वांग नुम व्यवायः तस्मिन् अट्कुप्वांग नुम व्यवाये। विचारयन्तु। सर्वैः व्याख्याकृद्भिः उक्तम् अणादि कर्तृक व्यवधानम् इत्युक्तम्। संक्षेपेण ब्रवीमि। अणादि कर्तृक व्यवधानम्, यदि अणादि कर्तृक व्यवधानम् तदा इदं व्याख्यानं विवरणं सर्वथा असंगतम्। यदि टीकाकृद्भिः उक्तं कथम असंगतम्, तदा कारणम् इदं व्यवायेति कृदन्त शब्दः। व्यवायेत्याकारकं यत् पदं तत् कृदन्त शब्दः। यदि कृदन्त प्रकृतिकः अयं शब्दः तदा कर्तुकर्मणोः कृति कृदन् योगे कृत् योगे अनुक्तं यत् कर्म अनुक्तश्च यः कर्ता तत्र षष्ठी भवति। यदि अट्कुप्वांग नुम्भिर्व्यवायः यदि कर्तरि तृतीया तदा कथमयं समासः भाष्यकृता कृतः अट्कुप्वांग नुम्भिरिति। अट्कुप्वांग नुमः व्यवायः अट्कुप्वांग नुम व्यवायः
केचन विद्वांसः एवं ब्रुवते, केचन विद्वांसः एवं वदन्ति, किम ते कथयन्ति, कर्तरि तृतीया नास्ति, ते कासिकेयाप्यासन् तेपि एवं प्रतिपादयन्ति अत्र कर्तरि तृतीया नास्ति। मया उक्तं भवद्भिः किम अनुभूतं तत्त्वम्, यदि कर्तरि तृतीया नास्ति षष्ठी तत्र न दृश्यते अनुम्भिर्व्यवायः भाष्यकृता उक्तं तर्हि तृतीया कस्मिन् अर्थे, तैरुच्यते कर्णे तृतीया। यदि कर्णे तृतीया तर्हि सर्वेपि टीकाकाराः असंगता सन्ति। सर्वैः टीकाकृतभिः एवं प्रतिपादितं किम अणादिकर्तृक व्यवधान विशिष्टम एवं प्रतिपादयन्ति टीकाकाराः। यदि अणादिकर्तृक व्यवधान विशिष्टम तर्हि भवतां मतानुसारम एवं स्यात् अणादिकर्णकम यद व्यवधानम इति स्यात्, किंतु अणादिकर्णकम एतादृशं व्याख्यानं केनापि नोक्तम् अणादिकर्तृकं व्यवधानं सर्वैरुक्तं कथं तृतीया भविष्यति कर्तरि कर्तुकर्मणोः कृतीति सूत्रं कथं न प्रवर्तते। भवतां वक्तव्यस्य निष्कर्षः वक्तव्यः। इदानीं नाहम् अधिकं वक्तुम् ईहे निष्कर्षं वदतु, चिन्ता नास्ति, निष्कर्षं वदतु। समयः अस्ति न? न निष्कर्षस्तु निमेषद्वये वक्तुं शक्यते। समयः निमेषद्वयमस्ति। हाँ, निमेषद्वये निष्कर्षः निष्कर्षमात्रं। कः निष्कर्षः भवतः? केवलं निष्कर्षं वदतु। तर्हि निष्कर्षस्तावत् अत्यन्तं गूढतमः। गूढतमस्यास्य निष्कर्षस्य निष्कासने आचार्याः कश्चन क्लेशो भविष्यति। अतः सर्वं मम बुद्धौ नैके निष्कर्षाः निहिताः सन्ति। तर्हि सर्वेभ्यः अहं प्रयच्छामि, यत् सर्वेभ्यः प्रयच्छामि सर्वे सावधाना भवेयुः। कथमिति चेत् कर्तुकर्मणोः कृतीति सूत्रम् अनित्यम्। तर्हि केवलं निष्कर्षं वदामि, अनित्यम्। यदि कर्तुकर्मणोः कृति इदं सूत्रम् अनित्यं तर्हि अनित्ये किं बीजम्? अत्रापि निष्कर्षः प्रदेयः। तो ही अनित्यमिदं सूत्रं तदा अनित्ये प्रमाणं तदर्हम् इति सूत्रम्। तदर्हम् इति सूत्रम्। अत्र तत्पदं कर्मबोधकम्। यथा विधिवत् इति पदम् आगतम्। विधिवत्, किं विधिवत् इति पदम् अत्र कथम् आगतम्? विधिम् अर्हति सूत्रं किमस्ति? तदर्हम्। तर्हि आचार्यैः उक्तं तत्पदं कर्मबोधकं द्वितीयान्तम् अर्हमिति कृदन्तबोधकं, तत्र तस्य अर्ह्यं तदर्हम् इति कथं नास्ति? यदि समासः तर्हि कथं भाष्यकारो ब्रूते अत्र पदद्वयम्? तदि तदर्हमिति कर्मबोधक पद निर्देशात् अस्माभिः कल्पते कर्तुकर्मणोः कृतीति सूत्रम् अनित्यम्। अनित्यत्वात् अट्कुप्वाङ् नुम्भ्यवाये इत्यत्र न प्रवर्तते। अतः अट्कुप्वाङ् नुम्भिर्व्यवायः इति भवति। एवं च आचार्य, इदानीम् अस्माकम् अग्रिमं सत्रं वर्तते, अपि च कश्चित् अहं कालः अन्येषां तत्र इदानीम् उपसंहरामि। बहुकालः मया गृहीतः, नैके सिद्धान्ताः उद्भाविताः। हस्यला इति सूत्रस्य उपरि सामीप्यं षष्ठ्यर्थः संभवति न वा इति नागेशस्य प्रतिज्ञावाक्यं। दीक्षितस्य सिद्धान्तभूतं वाक्यं सामीप्यं षष्ठ्यर्थः अनयोर्को भेदः इत्यस्मिन् विषये महती चर्चा मया कृता। किंच अभिधान विषये उद्भूत कर्म अनुद्भूत कर्म एतस्मिन् संदर्भे सामर्थ्यं कीदृशं, कथं सर्वैः अनुभूयते, कथं करोति तो उद्भूतं, कटक क्रियते अनुद्भूतम् एतस्मिन् विषये सर्वेपि संदर्भाः मयात्र उद्भाविताः। किंच नैके सिद्धान्ताः कतिपय सिद्धान्त इति संदर्भे गृहीताः सन्ति, किन्तु अल्पीयसा कालेन सर्वं मयात्र उपस्थापितम्।
केचन विलंबेन समागताः मन्येऽहं नैव श्रुताः अस्माकम् अत्यन्तं स्नेहभाजः अशोक कुमार मिश्र महाभागाः ईश नारायण द्विवेदी महाभागाः अम्बरीशाः एवं भूताः नैके विद्वांसः अत्र समागताः एते सर्वेपि काशीं उषित्वा अध्ययनं कृतवन्तः अनुदिनं तत्र षड्होरा पर्यन्तम् अद्यापि मया अध्यापते व्याकरण शास्त्रस्य सम्यक् अनुभवः अस्माभिः क्रियते एते सर्वेपि सिद्धान्ताः संक्षेपेण मया उपस्थापिताः दूरतः समागत्य मम मनसि आसीत् या तपस्या मया कृता यादृशं तपः मया आचरितं समग्रस्यापि तपः उद्भावनमत्र करिष्यामि तपसः उद्भावनमत्र करिष्यामि किन्तु समयः अल्पीयान् वर्तते अल्पीयसा कालेन यत्किमपि मम मनसि ममाभ्यासः मम च संकल्पः यादृशः अस्ति तत्सर्वं भवतां पुरतः मया उपस्थापितः अत्रैव अहं विरमामि सर्वेभ्यः तत्र नमः ये सन्ति ज्येष्ठाः तेषां कृते प्रणामाञ्जलयः ये सन्ति अस्माकं शिष्यभूताः तेभ्यः सर्वेभ्यः आशीर्वचांसि मया प्रदीयन्ते इत्येव उक्त्वा अहं विरमामि धन्यवादाः धन्यवादाः रमाकान्त पाण्डे महोदयेभ्यः किञ्च विदुषां सकाशे सम्प्रार्थ्यते यत् भवद्भिः उक्तः विषयः पुनः इतः परं वक्ष्यमाणश्च विषयः पत्ररूपेण दीयते चेत् अस्माभिः तत्र प्रकाशः क्रियते येन छात्रेण अत्युपयुक्ताः भवेयुः अतः कृपया सम्प्रार्थ्यन्ते कृपया पत्रमाध्यमेन भवद्भिः लेखः देयः इति अस्तु अग्रे भागवत शरण महोदयैः स्वविषयः उपस्थाप्यते पाणिनीय सूत्र प्रत्याख्यान समीक्षा इति विषयः कृपया 20 निमेषात्मके समये वक्तव्यांशः तत्र वक्तव्यः इति सम्प्रार्थ्यते तत्र बहवः प्रतीक्षमाणाः सन्ति अतः व्याख्या मुद्रां करसरसिजे पुस्तकं शंखचक्रे बिभ्रद् भिन्न स्फटिक रुचिरे पुंडरीके निषण्ण अमलान श्री रमृत विशदेरंशगत प्लावयन्माम् आविर्भूयाद् दनग महिमा मानसे वागधीश कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः एतस्याः परिषदः अध्यक्षाः आचार्याः ललित कुमार त्रिपाठी महाभागाः अस्माकम् अनुजकल्पाः आचार्याः रमाकान्त पाण्डेयाः आचार्याः देवदत्त शिंदे महाभागाः आचार्याः भारतभूषण त्रिपाठी महाभागाः आचार्याणां नाम दत्तात्रेय साधु नाम दत्तात्रेय महाभागाः आचार्याः कोराल् सुब्रह्मण्यं महाभागाः आचार्य मल्लाहार कुलकर्णी महाभागाः पंडित व्रजेन्द्र मिश्र महाभागाः आचार्याः मनोज मिश्र महाभागाः अन्ये समेपि सुरभारती समुपासकाः विद्वांसः विदुष्यश्च छात्राश्च अयं जनः व्याकरणशास्त्रस्य विद्यार्थी वर्तते अतः विद्यार्थी केवलं विद्यामेव वाञ्छति किमपि अन्यत्र तादृशश्रम तस्य न भवति महाभाष्ये कश्चन विचारः साम्प्रतं चलति एतस्य जनस्य अतः महाभाष्ये अनेके विचाराः समागताः भवन्तः जानन्ति यत् महाभाष्ये 10,000 सूत्राणि प्रत्याख्यातानि सन्ति प्रत्याख्यान विषये किं स्वरूपमस्ति कथं प्रत्याख्यानं भवति प्रत्याख्यान शब्दस्य किं तात्पर्यम् इति विषये किञ्चित् अयं जनः तत्र भवतां समक्षं किञ्चित् वक्तुं कामयते प्रत्याख्यान शब्दस्य तावत् वाचस्पत्यकोशे निराकरणम् इति अर्थः दत्ता वर्तते
एवं शब्दकल्पद्रुमे निराकरणं निरसनं प्रत्यादेशः निराकृतिः एते अर्थाः तत्र अमरकोशेऽपि कथिताः सन्ति प्रत्याख्यानं निरसनं प्रत्यादेशो निराकृतिः एवं रूपेण तत्र प्रत्याख्यान शब्द विषये अर्थाः दत्ताः सन्ति प्रत्याख्यान प्रत्याख्यायते इति प्रत्याख्यानं भावे लुटि सति प्रत्याख्यान शब्दः निष्पद्यते अथवा आख्यायते इति आख्यानं प्रतिगतम् आख्यानम् इति प्रत्याख्यानम् इत्यपि व्युत्पत्तिः कर्तुं शक्यते सामान्येन प्रत्याख्यान समये तत्र कात्यायनः महाभाष्यकारश्च कया रीत्या प्रत्याख्यानं कुरुतः इति विषये किञ्चित् स्थालिपुलाकन्यायेन विचारः करणीयः भवति यतोहि सूत्राणां प्रत्याख्यानम् एतौ एव कुर्वतः तत्र अन्ये केचन एतस्मिन् विषये न विचारयन्ति तत्र तावत् कात्यायनः यदा कस्यचित् सूत्रस्य प्रत्याख्यानं विदधाति अनारम्भो वा एवं रूपेण वदति यथा न धातुलोपार्धवति इति कथितं वर्तते एवमेव प्रयोग तत्र सूत्राणां प्रयोग निराकरण विषयेऽपि कथयति यदा दीधि वेविटाम् इति सूत्रे दीधिभ्योश्छन्दो विषयत्वात् दृष्टानुविधित्वात् च छन्दस्य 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 दीधे दधि दीधे दधि धयुः इति गुणदर्शनात् अप्रतिषेधः अप्रतिषेध इति कृतेन तत्र तस्य निराकरणं क्रियते सूत्रस्य एवं तदर्थं वर्तते एवमेव तत्र ज्ञापकात् अपि कथयति यथा बहुगुणपतुः संख्या इत्यादि सूत्र विषये अपि तत्र प्रत्याख्यानं विदधाति यद् बहुवादीनाम् अग्रहणं ज्ञापकात् सिद्धम् इति रूपेण एवं रूपेण कात्यायनस्य कथनं वर्तते एवमेव भाष्यकारः अपि तत्र कथयति तत्र एवं तत्र एकमत्र तत्र भिन्नरीत्या तत्र प्रदर्शनमिति प्रत्याख्यानं वदति नाजलो इति प्रत्याख्यान विषये तत्र सिद्धमनस्त्वात् इति ब्रूते कात्यायनः तस्य व्याख्यानं तत्र भाष्यकारः ईषद् विवृत यत् प्रयत्नमन्तस्थानां मत्वा सूत्रस्य प्रत्याख्यानं विदधाति इति चर्चा तत्र आसगता वर्तते एवं महाभाष्यकारः अयं योगः शक्यमकर्तुम् एवं रूपेण तत्र प्रत्याख्यानं विदधाति दीधिवेविटाम् इति सूत्रे तथा लिखितमस्ति एवमेव तत्र अनारंभो वा पुनरस्य योगस्य न्यायः एवं रूपेण न धातुलोपयार्धोतिके इति कथनं वर्तते न बहुव्रीहो इति गोनर्दीयस्त्वाः अकस्वरौ तु कर्तव्यौ प्रत्यङ्गं मुक्त संशयौ त्वत्कपितृको मत्कपितृ इत्ये भवितमिति पाठात् वा एतत्सिद्धम् इत्यादि विवेचनेन तत्र तहितश्चासर्विभक्ति कृण्वे जन्ताः क्तातो सुनकसुनः इति सूत्रत्रयं प्रत्याख्याति भाष्यकारः एवं रूपेण विचारः तत्र वर्तते अग्रे तत्र वदामि यतोहि एतत् प्रत्याख्यान विषये चर्चा एवमेव तत्र अन्यान्यानि सूत्राणि प्रत्याख्यातानि सन्ति येषां चर्चा कर्तुं न शक्यते समयाभावात् अतएव तेषां संख्या अस्माभिः कथिता वर्तते एतस्मिन् विषये विचारणीयं यत् प्रत्याख्यान विषये आचार्याणां मुख्या धारणा का विद्यते कां धारणामादाय तत्र आचार्याः कात्यायनः अथ च भाष्यकारः सूत्राणां प्रत्याख्यानं कुर्वन्ति तत्र पूर्वं कात्यायन विषये वदामः कात्यायनः तावत् सूत्र घटक वर्ण पदयोः उच्चारणं विनैव चेत् प्रयोगाः सिद्ध्यन्ति केनचित् उपाय विशेषेण तर्हि तदुच्चारणं न करणीयम् एवं मत्वा तत्र प्रत्याख्य किन्तु यदा तत्सूत्रादिकं विना कस्यापि तत्र प्रयोग सिद्धिः कथमपि न भवितुमर्हति चेत् तदा अवश्यं करणीयं भवति यथा अनेक मन्य पदार्थ इत्यनेन सिद्धे सत्यपि संख्या व्यासन्नादूराधिक संख्या संख्ये दिङ्नामानन्तराले तत्र तेन यदि स्वरूपे तेन सहेतुल योगे एतानि सूत्राणि न प्रत्याख्यायन्ते तेषां शेषात् विभाषा सूत्र प्राप्तस्य समासान्तक प्रत्ययस्य तेषाम् उदाहरणे वर्णाय तेषाम् आवश्यकता विद्यते इति प्रतिपादितं तत्र वार्तिकं वर्तते मत्वरथे वा पूर्वस्य योगस्य विधानात् कपभावार्थो वा इति वार्तिकद्वयेन तेषां सूत्राणां तत्र स्वीकरणं विदधाति कात्यायनः तेन ज्ञातं भवति यद् वार्तिकार उच्चारणकृत गौरवम् अधिकं मन्यते प्रतिपत्ति गौरवापेक्षया इति तात्पर्यं वर्तते महाभाष्यकारस्य प्रत्याख्यान विषये कं सिद्धान्तं मन्यते इत्यविवेचनीयमस्ति महाभाष्यकारः रेल्रिक्
इति सूत्र व्याख्यावसरे लृकारोपदेशस्य यानि प्रयोजनानि तत्र समुपन्यस्तानि तानि सर्वाणि निराकृत्य अन्ते कथयति रवत् प्रतिषेधाच्च इति वार्तिक व्याख्यानावसरे भाष्यकारः प्रतिपादयति रवत् प्रतिषेधाच्चैतत् सिद्ध्यति गुरोरवत इति वक्ष्यामि यदि अरवत इत्युच्यते होत्रीकारः अत्र न प्राप्नोति गुरोरवत ह्रस्वस्येति वक्ष्यामि स एव सूत्रभेदेन लृकारोदेशः पुलताद्यर्थासन् प्रत्याख्यायते सैषा महतो वंशस्तम्भाल्लट्वानुकृष्यते इति समाहितवान्। एतद् ग्रन्थस्य व्याख्यानं कुर्वन् कैयटः कथयति वार्तिककारस्य लृकार प्रत्याख्यानं निष्प्रयोजनम् इति वदति। एवमेव नागेशभट्टः कथयति यथा महतो वंशस्तम्भाल्लट्वानुकर्षणमयुक्तमेवं लृकार प्रत्याख्यानमिति गम्यते तदाह निष्प्रयोजनमिति सूत्रभेद परिकल्पनं विना क्लृप्त शिखे प्लुत साधनस्य अशक्यत्वात् निष्प्रयोजनमित्यर्थः। अनेन विवेचनेन सिद्धिति भाष्यकारः उच्चारण कृत गौरवापेक्षया प्रतिपत्ति कृत गौरवम् अधिकं मन्यते। अर्थात् तत्र बहुभिः तर्कैः युक्तभिः कदाचित् सूत्राणां तद्घटक वर्णपदानां वा प्रत्याख्यानं भवितुमर्हति, किन्तु सूत्र प्रत्याख्यान उच्चारण गौरवं प्रतिपत्ति गौरवापेक्षया अधिकं मत्वैव भवितुमर्हति, अन्यथा प्रत्याख्यानं न भवितुमर्हति कस्यचित् सूत्रस्य। महाभाष्यकारः अत्रत्य महाभाष्यग्रन्थेन प्रत्याख्यान विषयकं सिद्धान्तमत्रैवं रीत्या प्रदर्शितवान्। फलतः कुत्रापि अन्यत् प्रत्याख्यान विषये न किमपि अतिरिक्तं स्वविचारेण स्पष्टयति। अनेन लृकार सूत्र भाष्य प्रामाण्येन ज्ञायते यद् भाष्यकारः कस्यचिदपि सूत्रस्य प्रत्याख्यानं यत् प्रस्तौति तत् सम्मतं नास्ति, केवलं विचार प्रदर्शन रूपं वर्तते। इत्यस्मिन् विषये अग्रेपि वदामः। अतएव यमगणनम् इत्यत्र मकारानुबन्ध प्रत्याख्यानवसरेपि न किमपि समादधाति तत्स्वीकारपक्षे। महाभाष्यकारः भगवतः आचार्य पाणिनेर विषये महतीं श्रद्धां धारयति। अतएव वृद्धिरादि सूत्र भाष्ये स्वाभिप्रायं प्रस्तौति भाष्यकारः प्रमाणभूत आचार्यो दर्भपवित्रपाणिः शुचावकाशे प्राङ्मुख उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्राशक्यं वर्णेनाप्यनर्थकेन भवितव्यं किं पुनर्यथा सूत्रेण इति। एवमेव सूत्र भाष्येपि भाष्यकार तत्र पाणिनेः सूत्र विषये प्रतिपादयति भाष्यकारः नित्ये च यः शाकल भाक् समासे तदर्थमेतद् भगवांश्चकार सामर्थ्य योगान् हि किंचिदस्मिन् पश्यामि शास्त्रे यदनर्थकं स्यात्। संपूर्णे महाभाष्य व्याख्याने कैयटः प्रायः महाभाष्यकार वचनानि प्रत्याख्यान सूत्र विषये तथैव यथाभाष्यं व्याख्या स्वमतं न प्रस्तौति कुत्रापि, किन्तु तत्र सामर्थ्य योगादिति भाष्य ग्रंथं व्याचक्षाणः कथयति शास्त्र सामर्थ्यात् सूत्र व्याख्यानात् न किंचित पदमात्रमपीह अनर्थकमित्यर्थः इति कैयटस्य कथनं वर्तते। अत्र नागेश भट्टोपि तथैव प्रतिपादयति, कथयति स्वकीयां मुख्य धारणामत्र प्रस्तौति पदमात्रमपीति यत्र तु प्रत्याख्यायते तत्र स्पष्ट प्रतिपत्त्याद्येव प्रयोजनम् प्रत्याख्यानं तु तत्सामर्थ्याद्याश्रयणेन शुष्कतर्कैः विरुद्ध कल्पना करणाभावाय इति द्रष्टव्यम् एवं प्रयोजन कथनेपि बोध्यमिति भावः। अनेन भाष्य ग्रंथेन एतत् स्पष्टं भवति यत् सूत्राणां सूत्रघट वर्णपदानां वा प्रत्याख्यानं कात्यायनेन महाभाष्यकारेण वा तर्कैः सूत्रन्यासैः लौकिक प्रयोगैः तर्कद्वारा प्रयोजननिराकरणश्च क्रियते तत् केवलं भिन्न रीत्या विचार प्रदर्शन परमेव विद्यते, न तु तेषां दृष्ट प्रयोजन परकत्वं निरसन परकमस्ति। संभवति दृष्टफलगत्वे दृष्टफलकल्पनाय अन्यायत्वात् इति न्यायस्य जागरूकत्वात्। अतएव नागस भट्टोपि तत्र फलन्त्यं सूत्रे वक्ति सति संभवे दृष्टद्वारैव दृष्टद्वारैव अंगानाम् अदृष्टार्थत्वम् इति तदाशयः इत्युक्तवान् शेखरे।
वस्तुतस्तु उच्चारणकृत गौरवमेव गौरवं मन्यते न तु प्रतिपत्तिकृतं गौरवं गौरवं भवति इति न कश्चन सिद्धांत पूर्वसूरिभिः संस्थापितः। प्रतिपत्ति गौरवमपि तैः तथैव आद्रियते। अतएव शेखरे तत्र नागेशभट्टः प्रतिपादयति हलन्तमिति सूत्रे नहि वर्णाभिव्यक्ति जनक कंठाद्यभिघात गौरवमेव आदर्तव्यम न तु ज्ञान जनक मनोव्यापार गौरवमिति राजाज्ञास्ति। अर्थात सर्वेषु प्रत्याख्यातेषु सूत्रेषु सूत्र घटक वर्णपदेषु वा अयमेव सिद्धान्तो अंगीकरणीयः। यद्य प्रदत्त शुष्कतरकैः प्रत्याख्यानेन कंठताल्वाद्यभिघात कृत गौरवं भवति तथापि तेषां प्रत्याख्यानाय या महती प्रतिपत्तिः विधितर्कैः प्रदर्श्यते तया तदपेक्षया ज्ञानजनक मनोव्यापार रूपं यद् गौरवं तत्तु महद् गौरवं भवति। फलतः तेषां प्रत्याख्यानस्य अपेक्षया तत्स्वीकारे एव आवश्यकः इति स्वीकरणीयम्। सकल सूत्र वृत्तिकारः काशिकाकारः अपि उच्चारणकृत गौरवापेक्षया प्रतिपत्तिकृत गौरवम् अधिकं मन्यते। सः तत्र यमगणनमिति सूत्रभाष्ये सूत्रव्याख्याने कथयति केचित्तु सर्वाण्येतानि प्रत्याहार ग्रहणानि यकारेण भवन्तीति मकारानुबन्धं प्रत्याचक्षते तथा च सति गमह्रस्वादिति गमन नित्यम् इत्यत्रागमिनोर्झभोरभावादागमाभाव प्रतिपत्तौ प्रतिपत्ति गौरवं भवति इति काशिकाकारस्य कथनं वर्तते। एवमेव हरदत्तोऽपि एतस्मिन्नेव व्याख्याने कथयति यद्यागमिनोरभावस्तर्हि तत्र आगमिनः त्रयः आगमिनः पंचागमः वैषम्यात् संख्यानुदेशो न स्यात् नैष दोषः यथा संख्यम् इत्यत्र प्रमिति दशायां निर्देशगत संख्या साम्यम् आश्रीयते न त्वनुष्ठान समये प्रयोगतमिति चोद्य परिहारयोः क्रियमाणयोः प्रतिपत्ति गौरवं भवति इत्यर्थः। न्यासकारपि तथैव वदति अत्रैव। सः कथयति येषां तावत् आगमनागमिनः सन्ति तेषां यथा संख्यं भविष्यति झकार भकार तु पदान्तावगमिनौ न स्तः आगमोऽपि न भविष्यति इति पुनः परिहारो वाच्यः। एवं अनेक चोद्य परिहारेणागमिनोर्झभोरभावात् धेतोरागमाभाव प्रतिपत्तौ साध्यायां महाप्रतिपत्ति गौरवं भवेत्। तस्मात् पुनः तस्मादयुक्तं मकार प्रत्याख्यानमिति। अत्र महाभाष्यकारस्य तत्र एके महान्तः टीकाकारः सन्ति शिवरामेन्द्र सरस्वती महाभागाः। ते तत्र तेषां तत्र रत्नप्रकाशटीका वर्तते। तेऽपि तथैव कथयन्ति यमगणनानाम् इति सूत्रस्थ महाभाष्य ग्रन्थ व्याख्यावसरे यमन्ताड्डः इत्यत्र अयन्ताड्ड इत्युक्ते बाहुलकात् झकार भकारान्ताड्ड प्रत्ययो न भविष्यति इति न दोषः। तदेवं प्रतिपत्ति गौरवांगीकारेण अर्धमात्रालाघवेन मकारोनुबन्धः प्रत्याख्यातो भगवता भाष्यकृतः। सर्वज्ञ शिखामणेर्महादेवस्य तु मकारमनुबन्धतो अयमभिसन्धिः प्रतिपत्त्यर्थत्वात् शास्त्रस्य प्रतिपत्ति सौकर्यं यथा भवति तथैव किंचित् गौरवमप्याश्रित्य शास्त्रं प्रणेयम्। व्याख्यानतो विशेष प्रतिपत्ति नत्वगति गति अन्यथा प्रशोदरानि यथोपदिष्टम् इत्येतावदेव शास्त्रं स्यात्। एवं रूपेण प्रत्याख्यानं विदधाति तथैव न धातुलोप आर्धातुक धातुकम् इति सूत्र विषयेपि तत्प्रत्याख्यानं निराकरोति शिवरामेन्द्र सरस्वती। एवं अत्र सूत्र प्रत्याख्यान विषये तत्र भर्तृहरिः दीपिकायां भट्टो दीक्षित शब्दकौस्तवे एतौ तत्र यथा भाष्यं तथा ते एतौ तत्र व्याख्यानं कुर्वतः तथापि महाभाष्यसिद्धान्त एव यद्यनयोः सिद्धान्तस्तर्हि मन्ये एताववित्तया रीत्या प्रत्याख्यान सूत्राणां सिद्धान्ततः नाङ्गीकुरुता इति वक्तुं शक्यते। क्वचित् तु कैयटोपि महाभाष्यकृत व्याख्यान निराकरोति यथा उपसर्जनं पूर्वम् इत्यत्र। सः कथयति तत्र यदा उपसर्जनं पूर्वम् इत्यस्य प्रत्याख्यानं भवति तस्मिन् विषये कैयटः कथयति अबुध भ्रान्ति निराकारणायाश्रितमेव इत्यर्थः। इत्थं नागेश भिन्ना बहवो मनीषिणः नाङ्गीकुरु प्रत्याख्यानम्। एतस्मिन् विषये यद्यपि अधिकमपि
कथनीयं वर्तते, किन्तु मन्ये मम समयः सम्पूर्णः इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत। भागवत शरण महोदयेभ्यः धन्यवादाः समर्प्यन्ते। अग्रे भारत भूषण त्रिपाठी महोदयाः द्वितीया विभक्त्यर्थस्य वैविध्यम् इति विषये ध्येयं सदा परिभवघ्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चि नृतं शरण्यं भृत्यार्थियं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। मञ्चस्थाः परिसरनिदेशकाः, अस्य सत्रस्य अध्यक्षाः, परमश्रद्धेयाः प्रोफेसर ललित कुमार त्रिपाठी वर्याः, श्रद्धेयाः प्रोफेसर भगवत शरण शुक्ल महोदयाः, भाषितः समागताः श्रद्धेयाः प्रोफेसर रमाकांत पांड्ये वर्याः, उड़ीसातः समागताः श्रद्धेयाः दत्तात्रेय मूर्ति महोदयाः, श्रद्धेयाः डॉक्टर प्रियव्रत मिश्र महोदयाः, समक्षं राराज्यमानाः मुंबईतः समागताः प्रोफेसर मल्हार कुलकर्णी महोदयाः, श्रद्धेया विदुषी प्रोफेसर शिवानी महोदया, अन्ये अस्माकं बहिस्थात् समागताः श्रद्धेयाः आचार्याः, अस्माकं शोधच्छात्राः, भवद्भ्यः सर्वेभ्यः नमांसि समर्प्यन्ते। इदानीं प्रोफेसर रमाकांत पांड्ये महोदयैः, प्रोफेसर भगवत शुक्ल शरण महोदयैः अतीव गभीरं व्याख्यानम् अत्र प्रदायि। तत्र प्रोफेसर रमाकांत पांड्ये वर्येण उक्तं यत् कर्म द्विविधम् इति शेखरेण उक्तम्, उद्भूत कर्म अनुद्भूत कर्म। सर्वं कारकं द्विविधम्, कर्मपि द्विविधम्, अपादानमपि द्विविधम्, संप्रदानमपि द्विविधम्। कर्तुः भेदः वर्तते, परञ्च कर्तुः अपि द्वैविध्यम्। उद्भूतं कर्म अनुद्भूतं कर्म यथा तैः प्रत्यपानि, तथैव अपादानमपि उद्भूतम् अनुद्भूतं, संप्रदानमपि उद्भूतम् अनुद्भूतं। कथं ज्ञायते? यतोहि कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा विधीयते। तत्र
कर्म कर्तृवृत्ति व्यापार प्रयोज्य फलाश्रयत्वेनिच्छोद्यस्य कर्म संज्ञा भवति। यत्र एतादृशं कर्म न भवति, कुत्रचित् फलाश्रयस्तु वर्तते परंच इच्छोद्देश्यं नास्ति, तदर्थं पाणिनिना पृथक् सूत्रम् अनीप्सितं कर्तुरि तथा युक्तं चानीप्सितं। कुत्रचित् फलाश्रयः नास्ति, आधारः वर्तते, तत्रापि कर्मत्वेन तस्य प्रयोगः भवति। वस्तुतः अत्र लक्ष्यम् अनुसृत्यैव भगवता पाणिनिना सूत्रं व्यरचि। तत्र कश्चन तर्कः नास्ति यत् अत्र अयं नियमः प्रवर्तते तर्हि अत्रापि अस्मिन् वाक्येपि एष नियमः प्रवर्तेत इति कश्चन, यतोहि लक्ष्यं यादृशं तादृशं सूत्रं तैः कृतम्। अतः वैकुण्ठम् अधिशेते इत्यत्र आधारः वर्तते, तथापि तत्र वाक्यप्रयोगः तादृशः वर्तते। अतः आचार्यैः अधशीनस्थासां कर्म, अत्र कर्म आधारत्वं वर्तते, तत्र आधारत्वम् अनुद्भूतम्। यतोहि अनेन सूत्रेण कर्मसंज्ञा विधीयते, अतः आधारत्व समानाधिकरण कर्मत्वतः कर्म संज्ञां विधातुम् इदं सूत्रम् आचार्यैः विलेखि अधिशीनस्थासां कर्म। तथैव सूत्रं वर्तते दिवः कर्म च, करणस्य कर्मसंज्ञा विधीयते, तत्र करणत्व समानाधिकरण कर्मत्वतः कर्मसंज्ञां विधातुम् इदं सूत्रम्। अत्र करणत्वम् अनुद्भूतं, कर्म उद्भूतं। तथैव कथितञ्च इति सूत्रेण कर्मसंज्ञा विधीयते, गां दोग्धिपयः। तर्हि अत्र गवि अपादानत्वं वर्तते, तच्च अपादानत्वम् अनुद्भूतम्। कथितञ्च इति सूत्रेण तत्र यथा तैः उक्तं, वस्तुतः उद्भूतम् अनुद्भूतम् इति कथं ज्ञायते? शब्दशक्तिस्वभावात् तादृशः प्रयोगः दृश्यते। सप्त च ते ऋषयः इति उच्यते, तत्र संज्ञा न बुध्यते, किंच यदा सप्तर्षयः इति उच्यते तदा संज्ञा तत्र समायाति। तथैव शब्दशक्तिस्वभावः वर्तते, शब्दशक्तिस्वभावे प्रयोगः व्यवहारः नियामकः वर्तते, तादृशव्यवहारः वर्तते। तथैव कर्मसंज्ञा यत्र विधीयते तत्र तु द्वितीया भवति, अथ च तत्र द्वितीयार्थः विषयः वर्तते। द्वितीयार्थस्य वैविध्यं, तत्र द्वितीयायाः कर्म अर्थः। शक्तिः कारकं शक्तिमत् संक्षेपेण उच्यते, शक्तिः कारकं शक्तिमत् कारकम् इति पक्षद्वयं वर्तते। यदा कर्म द्वितीयार्थः तदा शाब्दबोधे मम प्रकृत्यर्थस्य कर्मणि अभेदेन अन्वयः भवति। ग्रामं गच्छति देवदत्तः, तर्हि देवदत्ता भिन्न कर्तृवृत्ति, ग्रामाभिन्न कर्मवृत्ति, संयोगानुकूल वर्तमानकालिको व्यापारः। यदा कर्मत्वं द्वितीयार्थः शक्तिः कारकं, तदा शाब्दबोधे भिन्नता समायाति। तत्र कर्मत्वं द्वितीयार्थः तदा प्रकृत्यर्थस्य निष्ठत्वसम्बन्धेन अन्वयो भवति। अथ च कर्मत्वस्य फले निरूपकतासम्बन्धेन अन्वयो भवति। कर्मवृत्ति अथवा ग्रामवृत्ति यत् कर्मत्वं तन्निरूपकं यः संयोगः, तथैव कर्तृत्वं यदि शक्तिः वर्तते, तृतीयार्थः कर्तृत्वं,
तदा शाब्दबोधे वैलक्षण्यम्। यदा कर्ता तृतीयार्थः तदा शाब्दबोधे वैलक्षण्यम्। अत्र एका इयं शरणिः शाब्दबोधस्य। इयं कारक विभक्तिः वर्तते, कारक द्वितीया विभक्तिः। तथैव उपपद विभक्तिः। वस्तुतः उपपद विभक्तिः अथ च कर्म प्रवचनीय युक्ते द्वितीया। अत्र आदौ कर्म संज्ञा विधि, कर्म प्रवचनीय संज्ञा विधीयते, ततः कर्म प्रवचनीय युक्ते इति सूत्रेण द्वितीया विधीयते। च कुत्रचित् साक्षात् द्वितीया विधीयते, यथा अभितः परितः समयानिकषाः प्रतियोगे द्वितीया। यत्र कर्म प्रवचनीय संज्ञाम् आश्रित्य द्वितीया विधीयते, तत्रापि द्वितीया उपपद विभक्ति वर्तते। तत्र द्वितीयायाः संबंधो अर्थः। यथा वृक्षं प्रति विद्योतते विद्युत्, अत्र लक्ष्य लक्षण भाव संबंधः। वृक्षं वृक्षं प्रति सिंचति इत्यत्र प्रति इत्यस्य लक्षणेक्थं भूताख्यान भाग वीप्सा, वीप्सा अर्थे प्रति इत्यस्य कर्म प्रवचनीय संज्ञा विधीयते। कर्म प्रवचनीय युक्ते द्वितीया इति सूत्रेण द्वितीया विधीयते। तत्र कर्म प्रवचनीय युक्ते द्वितीया, कुत्र द्वितीया स्यात्? तत्र संबंधस्य यो हि प्रतियोगिवाचकः शब्दः, तत्र द्वितीया विधीयते। अत्र वृक्षं वृक्षं प्रति विद्योतते विद्युत् इत्यत्र द्वितीयायाः अर्थः व्याप्य व्यापक भाव संबंधः। तर्हि वृक्ष विशिष्टं सेचनं वैशिष्ट्यंच व्याप्य व्यापक भाव संबंधेन, अथवा द्वितीयार्थः व्यापकत्वमिति उच्यते। तदा वृक्षनिष्ठया व्याप्यता, तादृश व्याप्यता निरूपिता या व्यापकता। अत्र वृक्ष पदार्थस्य निरूपितत्व संबंधेन द्वितीयार्थे व्यापकतायाम् अन्वयः। तर्हि वृक्षनिष्ठा या व्याप्यता, तादृश व्याप्यता निरूपिता या व्यापकता, तादृश व्यापकतावत् सेचनम्। तथैव यत्र यत्र विष्णुं प्रति लक्ष्मी, अत्रापि द्वितीया वर्तते। अत्र द्वितीयार्थः स्वस्वामी भाव संबंधः। तत्र विष्णु विशिष्टा लक्ष्मी वैशिष्ट्यंच स्वस्वामी भाव संबंधेन, अथवा स्वत्वं द्वितीयार्थः विष्णु निरूपिता यत् विष्णु निरूपितं यत् सत्वं तत्सत्ववती लक्ष्मी। तथैव कारक विभक्तावपि यत्र द्वितीया कारक विभक्ति भवति, तत्रापि द्वितीयायाः संबंधो अर्थः इति प्राच्यैः उक्तम्। यथा अकथितञ्च, प्राच्यैः तैः प्रत्यपादि अकथितञ्च इति सूत्रेण द्वितीया विधीयते। अत्र गाम्दोग्धिपयः, तर्हि प्राच्यैः उच्यते अत्र गाम् इत्यत्र गोपदोत्तर द्वितीयायाः सम्बन्धः अर्थः। कथं? यतोहि अत्र इयं द्वितीया षष्ठ्यपवादभूता। यदि अकथितञ्च इति सूत्रं न स्यात्, तदा अपादानत्वस्य अविवक्षायां का विभक्तिः स्यात्? तदा षष्ठी स्यात्। अतः अपादानत्वस्य अविवक्षायां शेषे षष्ठी इति सूत्रेण षष्ठी प्राप्यते, सा च षष्ठी संबंधे भवति। अतः अत्र
अपवाद भूता द्वितीया विभक्ति इत्यस्यापि संबंधो अर्थः। अतः द्वितीयायाः संबंधो कारक द्वितीयायाः संबंधो अर्थः प्राच्यानां मते। तर्हि मन्ये संबंधः व्यापकी भूतो अर्थः वर्तते। तर्हि वृक्ष गो संबंधी पयः कर्मकं दोहनम् इति प्राच्यानां। नव्यैः उच्यते यत् नहीं अत्र अपवादभूतत्वेनैव द्वितीयायाः सम्बन्धः अर्थः इति वक्तुं न शक्यते। यतोहि सर्वत्र सम्बन्धे षष्ठी प्राप्नोति, अथ च षष्ठीं सर्वत्र प्रबाध्य द्वितीयादि विभक्तिः विधीयते, तर्हि सर्वत्रैव सर्वासां विभक्तीनां सम्बन्धः अर्थः स्यात्। परञ्च प्राच्यैरपि सर्वत्र विभक्तेः सम्बन्धः अर्थः इति न स्वीक्रियते। अतः तैः नव्यैः उच्यते तथैव यथा सर्वत्र भवद्भिरपि न स्वीक्रियते तथा कर्म प्रवचनीय युक्ते द्वितीया कर्मणि द्वितीया अकथितञ्च इति सूत्रेण विधीयमाना या कर्मसंज्ञा तां कर्मसंज्ञाम् उद्दिश्य या द्वितीया विभक्तिः कर्मणि द्वितीया इति सूत्रेण विधीयते तस्याः द्वितीयायाः कर्म एव अर्थः। अतः गो कर्मकं पयः कर्मकं दोहनमिति। अष्टाध्याय्यां पाठसंरचनायां यो हि क्रमः वर्तते कर्मसंज्ञां कारकसंज्ञाम् आश्रित्य तत्र सर्वादौ प्राथम्येन अपादानसंज्ञा विहिता। तत्र अपादानसंज्ञा विधाने हेतुः वर्तते। अपादानम् उत्तराणि कारकाणि बाधन्ते। तत्र गाम्दोग्धिपयः इत्यत्र यदा तुः धातोः व्यापारद्वयार्थकवाचकः धू धातुः वर्तते तदा भाष्यकारैः उक्तं यत् अत्र फलाश्रयत्वेन गो इत्यस्य कर्मसंज्ञापि प्राप्नोति अथ च विभागाश्रयत्वेन गो इत्यस्य अपादानसंज्ञापि प्राप्नोति। उभयोः संज्ञयोः प्राप्तयोः का संज्ञा स्यात्? तर्हि पाठ संरचनाम् आश्रित्य आदौ अपादान संज्ञा वर्तते, अतः अपादानम् उत्तराणि कारकाणि बाधन्ते इति धिया अत्र अपादान संज्ञां कर्म संज्ञा बाधते, अतः तत्र द्वितीया भवति। तथैव सर्वत्र यथा देवदत्तः ग्रामं गच्छति, अत्र संयोगः वर्तते, व्यापारजन्यः यः संयोगः फलभूतः फलाश्रयस्य कर्मसंज्ञा विधीयते, तर्हि यथा देवदत्तः ग्रामं गच्छति इत्यत्र संयोगः ग्रामवृत्तिः वर्तते, तस्य संयोगाश्रयत्वात् कर्मसंज्ञा विधीयते, तथैव देवदत्तः अयमपि संयोगाश्रयः वर्तते, तस्यापि स्यात् कर्मसंज्ञा, अतः तत्रापि कर्तृसंज्ञा परा वर्तते, परत्वात् कर्तृसंज्ञा, तत्र क्रमः तादृशः वर्तते। कर्तृसंज्ञा अन्ते वर्तते, अपादान संज्ञा पश्चात् तत्र अपादान संज्ञा, ततः संप्रदान संज्ञा, करण संज्ञा, आधार संज्ञा, कर्म संज्ञा, ततः कर्तृ संज्ञा। संज्ञायाः क्रमे अस्ति तत्र वैशिष्ट्यम्, अतएव अपादान संज्ञां प्रबाध्य कर्म संज्ञा विधीयते तो हि परा वर्तते। तथैव आधारो अधिकरणम्, आधारस्य अधिकरण संज्ञा विधीयते। आधारः
कर्तृकर्म द्वारा फलाश्रयः कर्म भवति, व्यापाराश्रयः साक्षात् कर्ता भवति। तत्र कर्तृकर्म द्वारा यह व्यापाराश्रयः, कर्तृकर्म द्वारा यह फलाश्रयः, तस्य आधार संज्ञा विधीयते, अधिकरण संज्ञा विधीयते। तत्रापि उच्यते यदि साक्षात् आधारस्य कर्म साक्षात् आधारस्यैव अधिकरण संज्ञा स्यात्, तत्रापि एषा शरणिः यत् साक्षात् आधारस्य अधिकरण संज्ञापि प्राप्नोति, तथा यथा व्यापाराश्रयः साक्षात् व्यापाराश्रयस्य अधिकरण संज्ञा प्राप्नोति, अथ च व्यापाराश्रयत्वात् कर्तृसंज्ञापि प्राप्नोति, तत्रापि परत्वात् कर्तृसंज्ञा। तर्हि सूत्रक्रम सन्निवेशादेव यत् परत्व व्यवस्था वर्तते, अथवा यत्र पूर्वत्र सिद्धम् इति सूत्र व्यवस्था वर्तते, अथवा पूर्वपरिणित्यन्तराङ्गापवादानाम् उत्तरोत्तरं बलीयः, विप्रच्छेदे परम कार्यं विप्रच्छेदे अपरम कार्यम् इत्यादि यत् बाध्यबाधक भावः वर्तते, तत्र पाठ संरचना माध्यमेनैव एषा व्यवस्था उपपद्यते। समयः विषयः संक्षेपेण मया निरूपितः। पुनः उपस्थितान् सर्वान् प्रणम्य विरमामि। ओम। धन्यवादाः समर्प्यन्ते भारत भूषण त्रिपाठी वर्येभ्यः। अधुना दर्शनान्तरेषु पाणिनीय प्रभावः इति विषयम् अधिकृत्य प्रोफेसर दत्तात्रेय मूर्ति वर्याः वक्ष्यन्ति। सभायै नमः। श्रीगुरुभ्यो नमः। अत्र उपस्थितेभ्यः व्याकरणसिंहेभ्यः सर्वेभ्यः अपि नमस्कारान् समर्पयामि। 15 निमेषाः प्रदत्ताः वर्तन्ते। शास्त्रान्तरेषु पाणिनीयप्रभावः, तत्र कतिपय विशेषाः मया स्वीकृताः। तत्र प्रथमतः जनिकर्तुः प्रकृतिः, कर्तृकर्मणोः कृति, क्रियाविशेषणानां कर्मत्वम्, एवं न विभक्तो लक्षणा इत्येवं रूपेण वर्तन्ते। एकैकस्य विषयस्य 5 निमेषाः। तत्र जनुकर्तुः प्रकृतिः इति सूत्रं सिद्धान्तकौमुद्यां कारकप्रकरणे दरीदृश्यते। तत्र अनेन सूत्रेण पंचमी विभक्तिः विधीयते। जायमानस्य हेतुः अपादानसंज्ञा अनेन सूत्रेण विधीयते। ब्रह्मणः प्रजाः प्रजायन्ते इत्युदाहरणम्। तत्र जननं जनिः भावे इन् प्रत्ययः। तत्र मीमांसावार्तिककाराः एवं प्रत्यवतिष्ठन्ते। जनिः इति इक्स्तिपो धातुनिर्देशे इति इकानिर्देशः इति प्रथमः दोषः। तत्र जनिकर्तुः इत्यत्र जनेः कर्ता जनिकर्ता इत्यत्र समासः कथं युज्यते इति द्वितीयः दोषः। नाम तत्रापि पाणिनीयस्य प्रभावः एवं वर्तते इति। तर्हि दोषद्वयस्य समाधानम् अस्माभिः वक्तव्यम्। तृतीयः अंशः जनिकर्तुः प्रकृतिः, जायमानस्य हेतुः। हेतुशब्देन किं ग्राह्यम्? प्रकृतिः नाम उपादानकारणं वा निमित्तकारणं वा इति तत्र विचारः। तर्हि प्रथमदोषः कथं वारणीयः? इक्स्तिपो धातुनिर्देश इकानिर्देशः खलु। भवतु नाम को दोषः? यदि इकानिर्देशश्चेत् गम हन जन खन घसां लोपः किङ्गित्यनङ्गी इति सूत्रेण उपधालोपेन भाव्यम् इति एकः दोषः। तृजकाभ्यां कर्तरीति निषेधः अस्ति खलु। अतः जनेः कर्ता जनिकर्ता इत्यत्र कथं समासः भवति इति द्वितीयः दोषः।
अतः एते दोषाः वारणीयाः। अतएव जननं जनिः जनिघसिभ्याम् इन् इति सूत्रेण इन् प्रत्ययान्तः भवति, न तु इक् प्रत्ययान्तः। भवतु यदि इक् प्रत्ययान्तः भवति चेदपि दोषो वार्यते। तत्र शब्दरत्ने नागेशः एवं लिलेख गमेरिट् परस्मैपदेषु गमेः इति निर्देशात् कदाचित् लोपः भवितुं नार्हति। तत्र अन्यः अंशः वृद्धिः यदि इन् भावे इन् प्रत्ययः खलु तर्हि वृद्ध्या भाव्यं खलु इति। तर्हि अत्र वृद्धिः कुतो न भवति इति चेत् जनिवध्योश्च इति निषेधात् अतः वृद्धिः न भवति इति सूत्रविचारः। अत्र प्रकृतिशब्देन किं ग्राह्यम्, उपादानकारणं वा निमित्तकारणं वा इति चेत् काशिकादिषु पुत्रात् प्रमोदो जायते उदाहरणं वर्तते। अतः प्रमोदं प्रति पुत्रः निमित्तकारणं न तु उपादानकारणं। तर्हि प्रकृतिशब्देन किं ग्राह्यमिति चेत् उपादानकारणमेव ग्राह्यम् इति सर्वत्र वर्तन्ते। तर्हि पुत्रात् प्रमोदो जायते उदाहरणस्य का गतिः इति चेत् पुत्रे उपादानत्वम् आरोप्य कथंचित् तत् समर्थनीयम् इति तत्र लिखितं वर्तते। तर्हि प्रकृतिशब्देन उपादानस्यैव ग्रहणमित्यत्र किं विनिगमकम् इति चेत् प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् इति शाङ्करभाष्ये प्रकृतिशब्देन उपादानकारणं गृहीतमिति कृत्वा प्रकृतिशब्देन तदेव अत्र स्वीक्रियते इति सिद्धान्तः। अतएव यतो वा इमानि भूतानि जायन्ते इत्यत्रापि पञ्चमी अनेनैव सूत्रेण कर्तव्या इति लिखितं वर्तते। अयम् एकः विषयः। नाम किमर्थम् एवं पार्थक्येन विभज्य उच्यते इत्युक्ते छात्राणां कृते शोधः एवं भवतु इत्येतदर्थमिति मे मनीषा। द्वितीयः विषयः कर्तृकर्मणोः कृति इत्यत्र विचारः श्रीमन्तः आचार्याः अवाक्षुः तदेव अत्र किञ्चित् अनुद्यते। अनेन सूत्रेण कृद्योगे षष्ठी विहिता, कृष्णस्य कृतिः जगतः कर्ता कृष्णः इत्युदाहरणानि प्रसिद्धानि। तत्र शेखरे एवं झटिति प्रश्नः कृतः स्तोकं पाकः इत्यत्र षष्ठी कुतो न भवति। यत्र कर्म धात्वर्थे भेदेन अन्वेति तत्रैव षष्ठी प्रवर्तते इति समाहितञ्च। तदनुपदमेव नन्वेवं ददैर्धुक्कस्य मातृभ्यो धायैरामोदमुत्तमम् इत्यत्र षष्ठी कुतो न इति शङ्का प्रदर्शिता। तत्र धायशब्दः कृदन्तः तद्योगे कर्मणि आमोदशब्दात् षष्ठ्याभाव्यं खलु षष्ठी कुतो न दृश्यते इति चेत् नागेशेन समाधानान्तरमुक्तं तदनन्तरं पश्यामः। अत्र खण्डदेवाचार्याः भाट्टरहस्ये एवं वदन्ति कर्तृकर्मणोः कृति इति सूत्रम् अनित्यम्। आचार्याः अवाक्षुः अनित्यत्वे किं मानम् इति चेत् तदर्हम्। द्वितीयान्तात् अर्हति इत्यर्थे वतिप्रत्ययः विहितः विधिमर्हति विधिवत् पूज्यः। सूत्रे विद्यमानः अर्हशब्दः कृदन्तः नन्दिग्रहपचादिभ्यो लुण्यचः इति अच्प्रत्ययान्तः। अतः तद्योगे षष्ठ्याभाव्यं खलु तस्य अर्हमिति निर्देष्टव्ये तदर्हमिति निर्देशाज्ञायते कर्तृकर्मणोः पूर्ति इति सूत्रम् अनित्यम्। अस्तु, अनित्यमिति अङ्गीकुर्मः। अनित्यत्वे फलानि कानि इति आलोचनीयम्। प्रौढमनोरमायाम् उपदेशशब्दः भावघयन्तः आहोस्वित् करणघयन्तः इत्यत्र एवं श्रूयते पङ्क्तिः न ह्युपाधेरुपाधिर्भवति इति भाष्यकृता अवहेलनाच्च इति। तत्र अवहेलनशब्दः कृदन्तः तद्योगे षष्ठ्या भाष्यकृतः अवहेलनात् इति वक्तव्यं खलु। भाष्यकृता तृतीया दृश्यते, तस्य समाधानमुक्तम्। अतः शोधकार्यं कथं भवेत् नाम अपाणनीयं भवति इति अन्ते अस्माभिः लिख्यते। अनित्यत्वं प्रतिपादितमिति कृत्वा अनित्यत्वस्य फलानि पूर्वम् अन्वेषणीयानि। अतः तत्र षष्ठ्यभावः एकं फलम् इति।
द्वितीयं फलम् आचार्याः इदानीम् उक्तवन्तः अट्कुप्वाङ् नुम्यवायेपि इति। तृतीयं फलं दधैर्दुःखस्य मातृभ्यो धायैरामोदम् इत्यत्र षष्ट्यभावः इति फलत्रयं लब्धम्। भवतु अतः अङ्गीक्रियते इति चेत् अस्माकं तु परमं प्रमाणं भवति महाभाष्यम्। अतः महाभाष्ये कर्तृकर्मणोः कृति इति सूत्रस्य अनित्यत्वं न प्रतिपादितमिति कृत्वा अनित्यत्वं तु नैव स्वीक्रियते। एवं तत्र पदद्वयं वा समासः वा इत्येवं विचाराः सन्ति। एवं तत्र समर्थविभक्ति का तद्धितेषु सर्वत्रापि कस्मात् समर्थोत्पद कस्मात् प्रातिपदिकात् विभक्तिः स्यात् इत्यत्र समर्थनिर्देशः अपेक्षितः वर्तते, सा च शङ्कापि वर्तते। अतः एवं अनित्य कर्तृकर्मणोः कृति सूत्रस्य अनित्यत्वे फलानि एवम् आगतानि, अतः एवं वक्तुं शक्यते खलु इति चेत् एवं स्वीकर्तुं न शक्यते भाष्यानुक्तत्वात्। तर्हि नागेशमते कथं तत्र दोषः वारणीयः इति चेत् गृहीत्वा। अतः गृहीत्वा इत्यध्याहारः कर्तव्यः। अध्याहृते तु न लोकाव्ययनिष्ठाकलर्थतृणामि सूत्रेण अव्ययोगे षष्ठी निषिद्धा इति कृत्वा तत्र षष्ठी विभक्तिः वार्यते इति एकं समाधानम्। इतोपि विचाराः सन्ति, परन्तु तत्र मा शब्दिका वर्तते। कुतः मा शब्दं कुरु इति वक्तुं सा उद्युक्ता अस्ति इति कृत्वा द्वितीयः विषयः। तृतीयः विषयः, सर्वेपि आर्थिकांशाः प्रायः तद्धितेष्वेव उपलभ्यन्ते। तत्र अन्यतमः विषयः भवति क्रियाविशेषणानां कर्मत्वं क्लीबता च। तत्र तद्धितेषु प्राग्वहतीयप्रकरणे तत्प्रत्यनुपूर्वमीपलोमकूलमिति सूत्रं वर्तते। द्वितीयान्तात् अर्हतीत्यर्थे ठक् प्रत्ययः विहितः, प्रतीपं वर्तते प्रातीपिकः इति। तत्रैव दीक्षितः झटिति एवं लिखितवान् क्रियाविशेषणत्वात् द्वितीया इति। तस्य आशयः ऋतुधातुः अकर्मकः खलु, अकर्मकत्वात् कथं कर्मणा साकं सम्बन्धः इति प्रश्ने क्रियाविशेषणत्वात् द्वितीया इति लिखितवान्। अतः क्रियाविशेषणानां कर्मत्वम् इत्यस्य पाणिनिमहर्षेः सम्मतिः अस्ति इति ज्ञायते। कुतः इत्युक्ते अयं विचारः सर्वत्र पाणिनीये एकत्र नोपलभ्यते। इयं परिभाषा वा अनुशासनं वा इत्यत्र प्रमाणं नोपलभ्यते। परिभाषा इति श्रीरदेवकृतपरिभाषावृत्तौ उपलभ्यते, अनुशासनमिति बच्छाजा व्याख्याने उपलभ्यते। परन्तु कर्तुरीप्सितं कर्म इति सूत्रस्यैव अनुवादः इति एकत्र उपलभ्यते। तर्हि अयं न्यायः कुत्र प्रवर्तते? क्रियाविशेषणानां कर्मत्वं क्लीबता च इति वचनं कुत्र प्रवर्तते? नाम संशयबीजं किम् इति चेत् ऊर्ध्वधातोः अकर्मकत्वात् कथं कर्मणा साकं सम्बन्धः इति प्रश्नकरणेन अयं न्यायः सकर्मकधातुस्थले एव प्रवर्तते इति वक्तव्यं, न तु अकर्मकधातुस्थले इति। यदि एवं स्वीकुर्मश्चेत् कश्चन भाष्यविरोधः। तत्र हतशायिकाः शय्यन्ते इति उदाहरणं वर्तते सार्वधातिके यकु इति सूत्रे भाष्ये। हतानां शयनानि यादृशानि तत्सदृशानि क्रियन्ते देवदत्तादिभिः इति वर्तते। तत्र उद्योते शयनं शायिका क्रियाविशेषणत्वात् जस् इति लिखितवान् उद्योतकारः। उद्योतग्रन्थं विना अन्ये सर्वेपि व्याख्यातारः शयनं शायिका क्रियाविशेषणत्वात् जस् इति लिखितवन्तः। कथमत्र अर्थभेदः इति चेत् तर्हि अर्थभेदः एवम् उपवर्णनीयः। प्राचीनमते सकर्मक अकर्मक धातु विभागमन्तरा धातु सामान्ये इदं वचनं प्रवर्तते। नागेशमते तु सकर्मकेभ्यः धातुभ्य एव इदं वचनं प्रवर्तते इति नियमः अस्ति। अतएव क्रियाविशेषणत्वात् प्रथमा बहुवचनमिति, क्रियाविशेषणत्वात् द्वितीया बहुवचनमिति। परन्तु नागेश शिष्ययोः मध्येपि नास्ति ऐकमत्यं। कलाव्याख्याने क्रियाविशेषणत्वात् जस् इत्येव लिखति। अयम् एकः विषयः। तत्र मध्ये अवान्तरपूर्वपक्षी एवं पृच्छति, भोः
हतशायिकाश्चय्यन्ते इति प्रयोगः अपप्रयोगः तं स्वीकृत्य तत्र प्रथमा वा द्वितीया वा इति विचारः अयुक्तः खलु इति। कथं तस्य अयुक्तता इति चेत् अयं भावे प्रयोगः। कर्मणि प्रयोगे तिङ्गा अनूद्यमाना क्रिया सत्वभूता भवति, लिङ्गसङ्ख्यान्वययोग्यता भवति। भावे पुनः तिङ्गा अनूद्यमाना क्रिया असत्वभूता भवति इति कृत्वा कथं तत्र हतशायिका शय्यते इत्येव खलु वक्तव्यं, हतशायिका शय्यन्ते इति प्रयोगः कथम् इति चेत् अस्य प्रश्नस्य समाधानं भूषणे कौण्डभट्टः लिखितवान्। अत एव भाष्यकारप्रयोगात् कदाचित् भावे बहुवचनं भवत्येव इति। इतोपि वैयाकरणं विषये बहवः विषयाः सन्ति। तत्र खण्डदेवः कथं लिखति, अत्र कथं तन्मते वर्तते इति चेत् उभसर्वतसोः कार्या धिगुपर्यादिषु त्रिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति कारिका सुप्रसिद्धा अस्माकं सिद्धान्तकौमुद्यां वर्तते। ततो अन्यत्रापि दृश्यते इति श्लोकचतुर्थपादेन क्रियाविशेषणेभ्यः द्वितीया विधीयते। ततः प्रतिपदोक्तेभ्यः अन्येभ्यः सर्वेभ्यः शब्देभ्यः द्वितीया विभक्तिः भवति इति तन्मते एतावद्मात्रमेव वर्तते। व्युत्पत्तिवादे तावत् आतिदेशिकी परिभाषा, स्तोकं पचति मृदु पचति इत्यादि द्वितीया संपादनार्थम् एषा परिभाषा आतिदेशिकी परिभाषा। वस्तुतः सूक्ष्मदृष्ट्या परिशील्यमाने समेषां दार्शनिकानां मते अयं न्यायः वर्तते, परन्तु विशिष्य शाब्दिकानां मते किं फलम्, क्रियाविशेषणानां कर्मत्वम् इत्यङ्गीकारे किं फलमिति चेत् अस्य प्रश्नस्य समाधानं लघुशब्देन्दुशेखरे ओस्सुपीति सूत्रे वर्तते। सकृल्वौ क्रियाविशेषणत्वात् यण् इत्यस्ति। सकृल्लुनीति इत्यर्थे सकृल्वौ। येरनेकाचो संयोगपूर्वस्य इति सूत्रं वर्तते, ओस्सुपीति सूत्रं वर्तते। आभ्यां सूत्राभ्यां यणादेशः विहितः, परन्तु अयं यणादेशः न सार्वत्रिकः, गतिकारकेतरपूर्वपदस्य यण्णेष्यते इति वार्तिकसत्वात्। एवं स्थिते सकृल्वौ इत्यत्र सकृदिति नैव गतिः नापि कारकं, कथं तत्र यणादेशः भवितुमर्हति इति चेत् अतः क्रियाविशेषणानां वचन अङ्गीकारस्य इदमेव अपूर्वं फलं। सकृदिति क्रियाविशेषणं भवति, अतः वचनाङ्गीकारे इदम् अपूर्वं प्रयोजनं भवति इति एकं प्रयोजनं भवितुमर्हति। इतोपि विषयाः सन्ति, सा माम् असकृत् पश्यति। निमेष समापयामि। एतादृशं शाब्दिकमते समेषां मते इदं वचनं वर्तते, तद् वदामि। तर्हि अत्र किञ्चित् वदामि। कर्तुरीप्सितं कर्म इति सूत्रेण कर्म धात्वरदावच्छति फलशालित्वं कर्मत्वम्। उदाहरणं तण्डुलं पचति, तत्र धात्वरदावच्छति फलशालित्वात् कर्मत्वम् अस्ति इति कृत्वा तत्प्रयुक्ता द्वितीया वर्तते। एवं स्थिते स्तोकं पचति मृदु पचति इत्यस्ति, तत्र धात्वरतावच्छेद फलं नास्ति, अतः तत्र कथं कर्मत्वप्रयुक्ता द्वितीया प्रवर्तते इत्याशङ्कायां तत्र द्वितीया सम्पादनार्थम् इदं वचनमारब्धं क्रियाविशेषणानां कर्मत्वं क्लीबता च इति। परिभाषारूपम् आतिदेशिकी परिभाषा केषाम्? अस्माकं मध्ये तत्प्रत्यनुपूर्वं विफलोमकूलम् इति। अतः स्तोकं पचति मृदु पचति इत्यत्र द्वितीया सम्पादनार्थम् इदं वचनं सर्वैरपि अङ्गीक्रियते। न कथं भवति? तत्र एवं व्यवस्था कृता, धात्वर्थव्यापारान्वये प्रथमा, धात्वर्थफलान्वये द्वितीया इत्येवं रूपेण व्यवस्था कृता इति एकः विषयः। पाकः एतत् सर्वम् अस्माभिः भूषणसारेपि लिखितं वर्तते। वस्तुतः शास्त्रान्तरे पाणिनीयप्रभावः इत्युक्ते एकः ग्रन्थः भूषणसार एव।
अरुणाधिकरणं कर्तृधिकरणं जञ्जभ्यमानाधिकरणं बहूनि अधिकरणानि तत्र आरचितानि वर्तन्ते परन्तु स्तोकस्य पाकः इति न भवति तत्र वैद्यनाथपायगुण्डेन एतेन स्तोकस्य पाकः इति वदन्ति ते मान्याः इति तत् स्तोकस्य पाकः इति नैयायिकानां मते वर्तते एवम् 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 आचार्याः सा आह्वयति माम् अतः इतोपि एकम् उक्त्वा एवम् इतोपि विभक्तो लक्षणा तत्रापि शास्त्रान्तरे वर्तते घटं जानाति इत्यत्र कथं द्वितीया भवति इति विचारः जानाति इच्छति यतते एते त्रयः सविषयकधातवः व्यापारमात्रबोधकाः फलं कदापि नैव बोधयन्ति इति सिद्धान्तः तर्हि तत्र घटशब्दात् कथं द्वितीया प्रवर्तते इत्याशङ्कायां भट्टाचार्याः व्युत्पत्तिवादे द्वितीयायाः विषयत्वे आख्यातस्य आश्रयत्वे लक्षणा इत्युक्तवन्तः अतः सुविभक्तो लक्षणा अस्ति तेषां मतमस्ति अत्र खण्डदेवाचार्याः कथं लिखन्ति इति चेत् अत्र लक्षणाश्रयणं युज्यते वा न वा समाधानद्वयं वदन्ति युज्यते इति न युज्यते इति युज्यते इत्यत्र किं प्रमाणं तत्र महाभाष्यमेव परमप्रमाणत्वेन सूचितवन्तः सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङ्गां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति तत्र द्वेकयोर्द्विवचनेकवचने इत्यादीनि सूत्राणि नियमार्थानि इति स्थितिः वर्तते कुतः लोके पादाः मे सुकुमाराः अक्षीणी मे प्रदर्शनीयानि इति प्रयोगः श्रूयन्ते ते च प्रयोगाः असाधवः कुतः पादगतद्वित्वमादाय पादौ मे सुकुमारौ अक्षिणी मे प्रदर्शनीये इत्येव प्रयोक्तव्यं खलु लोके यथेच्छं तेषां प्रयोगः भवति अतः तेषां साधुत्वसम्पादनार्थं द्वेकयोर्द्विवचनेकवचने इत्यादीनि सूत्राणि नियमार्थानि इति अस्माकं शाब्दिकसिद्धान्तः तत्र खण्डदेवः किं ब्रवीति एतदर्थमनावश्यकं पादाः मे सुकुमाराः अक्षीणी मे प्रदर्शनीयानि इत्यप्रयोगाः समीचीनाः जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रमस्ति खलु अतः तेपि साधवः एव तत्प्रसंगे अयं विचारः वर्तते अत्र लक्षणाश्रयणं विभक्तो लक्षणाश्रयणं युज्यते वा न वा इत्युक्ते सुपां कर्मादयोऽप्यर्थाः संख्या चैव तथा तिङ्गां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा नाम शास्त्रेण ये अर्थाः बोधिताः कर्तृत्वं कर्मत्वं करणत्वं संप्रदानत्वं अपादानत्वं तत्र लक्षणाश्रयणं न युज्यते शास्त्रेण ये अर्थाः न बोधिताः प्रतियोगित्वं अनुयोगित्वं विषयत्वं तत्र लक्षणाश्रयणं स्वीकर्तुं शक्यते इति वदन् श्वासयम् एवं प्रकटितवान् वस्तुतस्तु नात्र लक्षणा अत्र तावतु लक्षणा स्वीकर्तव्या इत्यत्र परमं प्रमाणं महाभाष्यमेव प्रदर्शितवान् वस्तुतस्तु नात्र लक्षणा इत्यत्रापि महाभाष्यमेव प्रदर्शयति पाणिनीयं प्रदर्शयति प्रथमम् उदाहरणं व्यत्ययो बहुलं व्यत्ययः नाम उल्लङ्घ्य गमनम् एकस्याः विभक्तेः स्थाने अन्यस्याः विभक्तेः स्थानं ऋजवः सन्तु पन्थाः ऋजवः इति बहुवचनं पंथानः इति प्रयोक्तव्यसः स्थाने सु आदेशः प्रोक्तः यदि विभक्तो लक्षणा स्यात् इदमनावश्यकम् इति बहूनि उदाहरणानि इतोपि कर्तृकर्मणोः कृति इत्येव प्रदर्शितम् अनेन सूत्रेण कुर्द्योगे कर्तरि कर्मणि च षष्ठी विधीयते इदं सूत्रं मास्तु सामान्यसूत्रमे भवतु तेने तत्रैव लक्षणया कर्तरि कर्मणि च षष्ठी विभक्तिः सिद्ध्यति खलु एवं सिद्धे सति विभक्तो लक्षणाश्रयणं कर्तुं न युज्यते अतः घटं जानाति इत्यत्र कर्मत्वसम्पादनार्थं विभक्तो लक्षणाश्रयणं कर्तुं न शक्यते इति इतोपि एवं
नाम छात्राणां कृते एवम् इतोपि षष्ठ्यतसर्थप्रत्ययेन येनपा द्वितीया इति सूत्रे प्रत्ययग्रहणं नास्ति। प्रत्ययग्रहणाभावेपि यथा प्रत्ययस्य ग्रहणं भवति तद्वदेव षष्ठी अथसुचु इत्येव सूत्रयितुं शक्यते। एवं दिवः कर्म च तत्र चग्रहणं किमर्थमिति चेत् संज्ञयोः समावेशार्थं तत्र संज्ञयोः वा कार्ययोः वा इत्येवं रूपेण बहवः विचाराः वर्तन्ते। एवम् आनन्दमयाधिकरणे तत्र विकारार्थे मयट् वा प्राचुर्यार्थे मयट् वा इत्यत्र षट् सूत्राणि प्रस्तुतानि व्याख्याने। अपैदीक्षितेन्द्रैः न्यायरक्षामणिग्रन्थे षट् सूत्राणि प्रस्तुतानि। अतः एतेषु विषयेषु यदि शोधनं भवेत् समीचीनं भवति इति मे मतिः। एवम् इतोपि एकं विस्तृतं भूषणसारे अभेदैकत्वसङ्ख्यानिर्णयः वर्तते। दर्शनान्तरे कुत्रापि नोपलभ्यते। केवलं साहित्यशास्त्रे रसगङ्गाधरे तस्य प्रस्तावः वर्तते। उक्तञ्च वाक्यपदीयकृता यथौषधिरसाः सर्वे मधुन्याहितशक्तयः अविभागेन वर्तन्ते संख्या तां तादृशीं विदुः इति। नाम अभेदैकत्वसंख्या नैयायिकानां मते नास्ति, मीमांसकानां मते नास्ति, केवलं साहित्य अलङ्कारशास्त्रे वर्तते। एवञ्च तत्र अभेदैकत्वसंख्या कुतः स्वीकर्तव्या इति चेत् राज्ञः पुरुषः इति वाक्यं वर्तते, इति समासः वर्तते। राज्ञः पुरुषः इत्यत्र विभक्तिश्रवणमस्ति, परन्तु समासे सति राज्ञः राजपुरुषः इत्यत्र उपसर्जनपदार्थे संख्याभानं नास्ति। तत्र संख्याभानं कुतो नास्ति? तत्र विभक्तिः लुप्तः। तर्हि सर्वथा न भवति इति वक्तुं न शक्यते। कुतः? प्रातिपदिकं सत्वं भवति, अतः अवश्यं संख्यायोगेन भाव्यम्। अतः तत्र का संख्या भासते इति आशंकायां सैव संख्या अभेदैकत्वसंख्या इत्युक्ते विगलितसंख्या इति व्यवहारः। अतः एवं रूपेण ये कुतः इत्युक्ते मया तु मम कृते शोधपत्राणि थीसिस् बहूनि आगतानि ह्यः सायङ्कालेऽपि आसीत्। कारकविमर्शः इति एकं तुलनात्मकम् अध्ययनं दीक्षितनागेशयोः मतभेदः इत्युक्त्वा प्रौढमनोरमायाम् एवमस्ति, शेखरे एवमस्ति इत्येवं विलिख्य प्रेषितवन्तः। तत्तु वस्तुतः छात्राणां परीक्षा नास्ति, ममैव परीक्षा। किं कृत्वा अत्र प्रेषणीयम्? छात्रकल्याणं खलु, छात्रार्थं खलु वयम् अत्र स्मः, तर्हि कथम् अत्र भवति इति उक्त्वा मम एतादृशक्लेशाः अध्यापकस्य मास्तु, यः एवाल्युवेट् करोति तस्य मास्तु, तस्य कल्याणमपि भवद्भिः द्रष्टव्यम् इत्युक्त्वा एतादृश अवकाशं दत्तवद्भ्यः सर्वेभ्यः नमस्कारान् समर्प्य अग्रिमं सत्रमपि अस्माकं वर्तते, अतः अहं क्षन्तव्यः अत्र उपविष्टैः विद्वद्भिरपि भवद्भिरपि। उत्तमम्। इदानीम् अल्पे समये एव वक्तव्यांशः सुष्ठु प्रतिपादितः प्रोफेसर् दत्तात्रेयमूर्ति महाभागैः, तेषां कृते धन्यवादाः समर्प्यन्ते। अग्रे डॉक्टर प्रियव्रत महोदयाः पाणिनीय धात्वन्तर निर्देशस्य भाषा वैज्ञानिकं समीक्षणम् इति विषयम् अधिकृत्य वक्ष्यन्ति। अत्र इदानीम् अग्रिमं सत्रं 11:50 खलु, अतः तद् आन्लैन् अपि प्रेजेण्टेशन् भवति, डेमो। हा, अच्छा, अस्तु अस्तु। तर्हि तद् किञ्चित् 5 निमेषपर्यन्तम् अग्रे नेतुं शक्यते वा? अस्तु, तर्हि 15 निमेषपर्यन्तं भवतां भाषणं भवतु। तावकं सर्वं पाणिनिबद्धमित्यधिगतं येनादुतीयोऽसि च यन्माहात्म्यवशादुदेति च परा वाक् वाच्यवैचित्र्यसूः तन्मे संविधि सामरस्य मधुना पुष्णातु लोकोत्तरं कलयतु कुशलं नः कोऽपि कारुण्यराशिः। नमः सदसे सदसस्पते नमो नमः। अधिवेदि बिभ्राजमानेभ्यः विद्वन्मचर्चिकाभ्यः गुरुकल्पेभ्यः समेभ्योऽपि नमो वाकं प्रशास्य अभिवेदि विभ्राजमानेभ्यः स्वस्वशास्त्रेषु कृतश्रमेभ्यः समेभ्योऽपि विद्वन्मतल्लिकाभ्यः नतिततीः समर्प्य यथामति यथा कालम् अनुसन्धानपरकम् एकं शोधपत्रम् अत्र प्रतुष्टुषामि। पाणिनीय धात्वन्तर निर्देशस्य भाषावैज्ञानिकं
समीक्षणमिति। तत्र बहवः धातवः धात्वन्तर निर्देशाः कृताः, यथा अस्थाने भू आदेशः, घ्रास्थाने जिघ्रादेशः। तेषां धात्वन्तर निर्देशानाम् अष्टाध्यायीक्रमे कथंकारं भाषावैज्ञानिकं विश्लेषणं कर्तुं शक्यते इति अनुसन्धानपरकदृष्टिः काचित् मदीया। कियत् तद् साफल्यं भजते इति विद्वांसः एव अत्र प्रमाणम्। लघुना उपायेन महान्तं शब्दसंसारं स्व उरसि धारयत् पाणिनीयं व्याकरणं नितरां चमत्करोति चित्तं शब्दजालचिन्तनपरायणानां। तत्र बहुभिः उपायैः निर्दुष्टशब्दान्वाख्यानं सहजेन सरलया रीत्या प्रतिपादितं महर्षिणा। उपायेषु तेषु धात्वन्तरख्यापनमिति कश्चन उपायविशेषः प्रकल्पितः, यथा घ्राधातोः जिघ्रादेशः, पाधातोः पिबादेशः इति। आर्षवाङ्मये पाणिनीयव्याकरणे च प्रयुक्तापि केचन धातवः पाणिनेः सूत्रविषयाः न भवन्ति। तेषामेव साधुत्वाय अत्र धात्वन्तरसाधनं क्रियते। अतो अत्र धात्वन्तरस्वरूपप्रदर्शनपूर्वकं धात्वन्तरसाधनं सभेदं सप्रमाणं च प्रस्तूयते। यस्य धातुर्निष्पत्ति केनचित् अन्येन समानार्थकधातुना प्रदर्श्यते सः धातुः धात्वन्तरं भवति। पुरा घ्रा जिघ्र इति समानार्थकं धातुद्वयं लोकविदितम् आसीत्। कालान्तरे अनयोः जिघ्र इति धातुर्लुप्तप्रायो अभवत्। अतः पाणिनिः स्वधातुपाठे घ्रा इति धातुं पठति, जिघ्र इति धातुं च तद् आदेशरूपेण निर्दिशति। अत्र आदेशरूप जिघ्र धातुः धात्वन्तरम्। इदं धात्वन्तरसाधनं कथम् इति प्रमाणम् अहं काशिका भरदत्त ग्रन्थेषु कथम् इति किञ्चित् प्रमाणम् अत्र संगृहीतवान्। इदं धात्वन्तरसाधनं सर्वादेशेन वर्णादेशेन आगमेन वर्णलोपेन वर्णविपर्ययेण स्वार्थिकप्रत्यययोगेन च सम्पाद्यते। आदौ क्रमशः बिन्दुशः अत्र विवक्ष्यामि। सर्वादेशेन धात्वन्तरसाधनं। सर्वादेशेन निष्पन्नाः धातवः धात्वन्तराणि भवन्ति। अत्र कञ्चित् प्रत्ययमाश्रित्य कस्यचित् धातोः स्थाने सर्वादेशो विधीयते। डॉक्टर रमाशंकर भट्टाचार्यः, डॉक्टर मंगलदेव शास्त्री, पातंजल महाभाष्यञ्च सर्वादेश रूप धातून् धात्वन्तर रूपेण स्वीकुर्वन्ति। भट्टाचार्य मतानुसारेण आर्धधातुक प्रत्यय विषये येषां सर्वादेशानां विधानम् उपलभ्यते ते सर्वे स्वतंत्र धातवः सन्ति। पाणिनिना तु प्रक्रियालाघवाय एव ते स्थान्यादेश भावेन कल्पिताः। डॉक्टर मंगलदेव शास्त्री महोदयोपि अस्तेर्भू भ्रुवो वचिः इत्यादि सूत्रे विधीयमान आदेशान् स्वतंत्र धातुरूपेण कल्पयति। तन्मते पुरा अस भुवि भूसत्तायाम् इति उभयविध धातुसत्ता आसीत्। तयोश्च सर्वलकारेषु प्रयोगाः भवन्ति स्म। कालान्तरे अस् धातु प्रयोगः आर्धधातुके लुप्तो अभवत्। तत्स्थाने च तत्समानार्थको भूधातुः प्रयुक्तो अभवत्। अतः केवलं शोधदृष्टि एव। अतः पाणिनिना आर्धधातुके अस्तेः भूरादेशं विधाय अयं लोकव्यवहारः प्रदर्शितः। भ्रुवो वचिः इति पाणिनिसूत्रविषयेपि तस्य इदमेव मतम्। पतञ्जलिरपि आदेशं शब्दान्तरत्वेन निर्दिशति। अत एव उक्तं तेन दाधाघ्वदाब् इति सूत्रव्याख्याने अथ युक्तं यन्नित्येषु शब्देषु आदेशाः स्युः बाढं युक्तं शब्दान्तरे इह भवितव्यं। तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिर्युक्ता इति। कालप्रवाहे केषाञ्चित् धातूनां प्रयोगः केषुचित् प्रत्ययेषु पुरुषेषु वचनेषु च लुप्तो अभवत् इत्यत्र कानिचित् प्रमाणान्यपि लभ्यन्ते। न्यासपदमञ्जर्यादीनां मतेन भक्षणार्थक अदधातुः लुङि सनि च प्रयुज्यते न प्रयुज्यते। अदनार्थको घस् धातुः आशिषि लिङि न प्रयुज्यते। व्यक्तवाग् अर्थको ब्रू धातुः आर्धधातुके न प्रयुज्यते। भट्टोजि दीक्षित मतेन प्रकथनार्थकः ख्या धातुः आर्धधातुके न प्रयुज्यते। परिभाषणार्थको वच धातुः कस्यचिन्मतेन अन्तिपरो न प्रयुज्यते, कस्यचिन्मतेन बहुवचने न प्रयुज्यते, कस्यचिन्मतेन झीपरे न प्रयुज्यते। पाणिनीयं व्याकरणम् अदेर्घस्लादेशं जग्ध्यादेशं च व्ययो वैरादेशं हन्तेर्वधादेशं अस्तेः भूरादेशं ब्रुवतेः वच्यादेशं आहादेशं च चक्षिणः ख्यायादेशं अजेर्विभावं श्रातेः श्रुभावं प्यायः पीभावं चायः कीभावं ह्रोः जिघ्रादेशं धमोः धमादेशं
सर्तेश्च धावादेशं निर्दिशति। एते आदेशाः सर्वादेशाः धात्वन्तराणि भवन्ति। घस्लादेशेन जग्ध्यादेशेन च धात्वन्तर साधनम्। लुंसनोर घस्लु घयपोश्च बहुलं छन्दसि लिट्यन्यतरस्यामिति सूत्राणि घस्लुर्भावे अचि उपसंख्यानमिति वार्तिकं च लुङादि प्रत्ययेषु अद भक्षणे इति स्थाने घस्लादेशं निर्दिशन्ति। तेन अघसत् जिघत्सति घासः प्रघसः घस्तान् नूनं जघास प्रघसः इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो घस्लादेशः धात्वन्तरम्। पाणिनिः गणपाठे अदभक्षणे घस्लृ अदने इति उभयविधं समानार्थक धातुं पठति। अयं गणपाठो घस्लृ धातोः स्वतंत्र सत्तां प्रदर्शयति। अद्मरः घस्मरः इत्यत्र तच्छिलादि कर्तृषु अद घस धातुभ्यां खमरच इति प्रत्ययो विधीयते। सृघस्यधः खमरच इति सूत्रेण घसेर् यत् खमरच प्रत्ययो विधीयते तदप्यस्य प्रकृत्यन्तरत्वं प्रमाणयति। जिनेन्द्र बुद्धिमतेन घस् धातुः प्रकृत्यन्तरमेव घस्लादेश विधानञ्च ज्ञापकम्। तदुक्तं न्यासे ननु च घस्लृ अदे अदने इत्येतस्य जघास जक्षतुः जक्षुः इति भविष्यति। अद भक्षणे इत्यस्य आद आदतुः आदुः अस्ति घसिः प्रकृत्यन्तरम्। सृगस्यदः क्मरच् इत्यत्र क्मरच् विधानात्। तत् कथमिह लिटि विकल्प विधानं घसे एतत् जिनेन्द्र बुद्धिमतम्। तत् कथम इह लिटि विकल्प विधानं घसेः प्रकृत्यन्तरस्य असर्व विषयत्व ज्ञापनार्थं। तेन तस्य सार्वधातुक आर्धधातुके च यत्र लिंगं नास्ति वचनं च तत्र प्रयोगो न भवति। हरदत्तोपि पूर्वोक्तमतं समर्थयते। तदुक्तं पदमञ्जर्यां ननु सृघस्यदः क्मरच् इति वचनात् घसिः प्रकृत्यन्तरमस्ति। सत्यम् अदेः आत्सीत् अत्सिषति अनिष्टं रूपं मा भूत् इति योगारंभः इति। हरदत्तमतेन शपि परस्मैपदे लिटि वलादौ अर्धधातुके क्मरचि च घसेः प्रयोगो भवति। आशिषि च अस्य अप्रयोगः। तदुक्तं पदमञ्जर्यां प्रकृत्यन्तरस्य असर्व विषयत्व ज्ञापनार्थमिदं। तेन यत्र लिंगं वचनं वा नास्ति तत्र तस्य प्रयोगो न भवति। तत्र लृदित्करणं लुङि प्रयोगस्य लिंगं घसिश्च सान्तेषु इति अनुदात्त पाठो बलादौ आर्धधातुके सृघस्यधः क्मरच् इति वचनं क्मरचि भुवादौ परस्मैपदिषु पाठात् परस्मैपदे प्रयोगः इति। तदेवं घसेः प्रकृत्यन्तरत्वं पाणिनीयं सूत्रं गणपाठः न्यासवचनं पदमञ्जरि वचनं च प्रमाणम्। अत्र वयादेशेन धात्वन्तर साधनं वेयो वैः इति सूत्रं लिटिपरतो विकल्पेन वेयो वयादेशं निर्दिशति। तेन उवाय उवैथ उवय इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो वयादेशो धात्वन्तरम्। ग्रहिज्या वैव्यधि लिटि वैयो इति सूत्रयोः निर्दिष्टो वयधातुः एव अस्य धात्वन्तरत्वे प्रमाणम्। वयादेशस्य धात्वन्तरत्वाद् वयादेश विधायक सूत्रस्य अयमेव अर्थः कार्यः। वेयो वै वेयः स्थाने विधीयमान वयादेशो धात्वन्तरम् तच्च लिटि विकल्पेन प्रयुज्यत इति। एवं वधादेशेन धात्वन्तर साधनं हनो वध लिङि लुङि च आत्मनेपदेषु अन्यतरस्यां हनश्च वधः इति सूत्राणि हनो वा यद् वधश्च वक्तव्यः इति वार्तिकं च लिङादि प्रत्ययेषु हन्तिर्वधादेशं निर्दिशन्ति। तेन वध्यात् अवधीत् अवधिष्ठ वधश्चौराणां वध्य इति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानो वधादेशो धात्वन्तरम्। पाणिनीयं सूत्रं काशिकावृत्तिः हरदत्तः दीक्षिता हेमगणि प्रभृतयः वैयाकरणाश्च स्वतंत्र वधधातुमेव स्वीकुर्वन्ति। जनिबध्योश्च इति सूत्रे पाणिनिना वधधातुः स्वतंत्र वधधातु रूपेण पठितः। काशिकाकारोपि तथैव अंगीकुरुते। तदुक्तं काशिकावृत्तौ वधिः प्रकृत्यन्तरं व्यञ्जनान्तोऽस्ति तस्य अयं प्रतिषेधो विधीयते। भक्षकश्चेन्न विद्यते वधकोऽपि न विद्यते इति हि प्रयोगो दृश्यते। भूभावेन धात्वन्तर साधनम् इति एकं तेगा हम किञ्चित् शॉर्ट करोमि। वचादेशेन आहादेशेन च धात्वन्तर साधनम्। ब्रुवो वचिः इति सूत्रम् आर्धधातुक विषये ब्रुवेर्वचादेशं निर्दिशति। तेन वक्ता वक्तुं वक्तव्यम् इति प्रयोगाः निष्पद्यन्ते। अत्र वचिः आदेशो धात्वन्तरम्। धातुपाठे ब्रूयः व्यक्तायां वाचि
वच परिभाषणे इति उभयविधः समानार्थको धातुः उपलभ्यते। अयं धातुपाठ एव वच्यादेशस्य धात्वन्तरत्वं प्रमाणयति। भ्रुवो वचिः इति सूत्रानुसारेण आर्धधातुके सर्वत्र भ्रूधातु स्थाने वचेः प्रयोगः आवश्यकः, परञ्च कुमारिलकृते तन्त्रवार्तिके उद्धृते व्रमणात् इति पदे आर्धधातुकेपि नायं वचिः आदेशो दृश्यते। व्रमणात् इति पदं ल्युट् प्रत्ययान्तं कुमारिलभट्टः पदमिदं साधु मन्यते। अतएव उक्तं तेन तन्त्रवार्तिके कार्त्स्न्येऽपि व्याकरणस्य निरुक्ते हीनलक्षणा बहवो यद् ब्राह्मणो व्रवणात् इति भ्रुवो वचिरिति वच्यादेशमकृत्वेव व्रवणात् इत्युक्तम्। तदेव अयं वचिरादेशो यत् स्वप्रवृत्तियोग्यस्थलेऽपि न प्रवर्तते तदेव अस्य धात्वन्तरत्वे प्रमाणम्। किञ्चित् इतोपि शार्ट् करोमि। ख्यायादेशेन धात्वन्तर साधनं चक्षिणः यतोहि आचार्याणां निर्देशः 15 निमेषेषु एव, अतः किञ्चित् ख्यायादेशेन धात्वन्तर साधनम् इति कानिचन उदाहरणानि सङ्गृहीतानि सन्ति। ख्यायादेशेन धात्वन्तर साधनं चक्षिणः ख्याय इति सूत्रम् आर्धधातुके चक्षिणः ख्यायादेशं निर्दिशति। तेन आख्याता आख्यातुम् आख्यातव्यमिति प्रयोगाः निष्पद्यन्ते। अत्र विधीयमानः ख्यायादेशः धात्वन्तरम्। चक्षिणः ख्याय इति सूत्रानुसारेण आर्धधातुके सर्वत्र चक्षिणः ख्यायादेशेन भाव्यम्, परञ्च दुर्जनाः संचक्ष्याः विचक्षणः पंडितः नृचक्षा राक्षसा इत्यत्र ण्यत् अन अस् इति आर्धधातुक प्रत्ययेषुपि नायं ख्यायादेशो दृश्यते। यदयं ख्यायादेशः स्वप्रवृत्तियोग्य स्थलेऽपि न प्रवर्तते तदेव तस्य धात्वन्तरत्वे प्रमाणम्। वार्तिककारस्तु वर्जने प्रतिषेधो वक्तव्यः असनयोश्च प्रतिषेधो वक्तव्यः इति वार्तिकाभ्यां पूर्वोक्त प्रयोगान् साधयति। न्यासकारो न ध्याख्या प्रूमूर्च्छिमदाम् इति सूत्रपठित ख्या धातुना ख्या ख्या इति उभयविध धातुर्ग्रहणं करोति। तथा हि न्यासः ख्या प्रकथने चक्षिणः ख्याय इति च द्वयोरपि ग्रहणम् इति। न्यासकारस्य इदं व्याख्यानं ख्याख्ययोः ऐक्यं दर्शयति, येन चक्षिणः ख्यायादेशस्य धात्वन्तरं सिद्ध्यति। विभावेन धात्वन्तर साधनम् अजेर्व्यघयपोः इति सूत्रं घयपं च वर्जयित्वा आर्धधातुके अजेर् विभावं निर्दिशति। अजिर इत्यत्र अजिर शिशिर शिथिर इति औणादि सूत्रेण अजधातोः किरच् प्रत्ययो निपात्यते। अयं किरच् प्रत्ययः आर्धधातुकः। अत्र आर्धधातुकेऽपि नायं विभावो दृश्यते। यदयं विभावः क्वचित् स्वप्रवृत्तियोग्य स्थलेऽपि न प्रवर्तते तदेव अस्य धात्वन्तरत्वे प्रमाणम्। भाष्येण काशिकया च संज्ञायां बाहुलकेन विभावः कल्प्यते। अत्र प्रमाणं बहुलं तणि इति भाष्यवचनं संज्ञा छन्दसो इति वक्तव्यमिति काशिकावचनं च। विभावस्य धात्वन्तरत्वे अजेर्व्यघयपो इति सूत्रस्य अयमेर् अर्थः कर्तव्य। अजेर्विधीयमानो विभावो धात्वन्तरं तच्च आर्धधातुके प्रयुज्यत इति। श्रुभावेन धात्वन्तर साधनम् इतोपि उदाहरणद्वयं दत्वा अहं विरमामि। श्रुभावेन धात्वन्तर साधनं श्रुतं पाके इति सूत्रेण तप्रत्यये परतः पाकार्थे श्राधातु स्थाने विकल्पेन श्रुभावो निपात्यते, परञ्च अयं श्रुभावो न सर्वत्र तप्रत्यये विकल्पेन लभ्यते। अयं श्रुभावः क्वचित् नित्यत्वेन लभ्यते, क्वचित् च सर्वथा तदभावो दृश्यते। श्रुतं क्षीरं श्रुतं हविः इत्यत्र नित्यमेव श्रुभावो दृश्यते। श्राणा यवागुः इत्यत्र च सर्वथा तदभावः। सूत्रार्थ विरुद्धा एते प्रयोगाः श्राद्धातोः श्रुभावस्य धात्वन्तरत्वं प्रकल्पयन्ति। पी भावेन धात्वन्तरमिति, एवं जिघ्रादेशस्य धात्वन्तरमिति, धमादेशस्य धात्वन्तरमिति, धावादेशस्य धात्वन्तरमिति, वर्णादेशेनापि धात्वन्तरत्वं साध्यते, वर्णविपर्ययेणापि धात्वन्तरत्वं साध्यते, स्वार्थिकप्रत्यययोगेनापि धात्वन्तरत्वं साध्यते इति एतावत् समासेन संक्षेपेण कानिचन उदाहरणानि अत्र प्रस्तूय मह्यम् एतादृश वैयाकरण मूर्धन्यानां मध्ये अवसरं कल्पितवद्भ्यः समेभ्योऽपि शास्त्रमचर्चिकाभ्यः नमो वाकं प्रशास्य विस्तराद् विरम्रमीमि। धातु धातु पूर्वम
तेन ऋक् रि इत्यत्र आगमेन संकेत्यते यत् आसीत् पूर्वं द्राधातुः, द्राधातुः पश्चात् दरिद्रधातुः। एवं सति सामाजिक अर्थविस्तारोऽपि ज्ञातो भवति। यो अस्ति यो यः वस्तुतः निद्राति स एव अन्ते पश्चात् कालिके दरिद्राति इति भाव्यम्। धन्यवादः। सप्रमाणं धात्वन्तर निर्देशः इति कश्चन विशिष्टः विषयः प्रस्तुतः प्रियव्रतमिश्र महोदयैः। तेभ्यः कार्यक्रमपक्षतः धन्यवादाः समर्प्यन्ते। अधुना अध्यक्षभाषणं कुर्वन्तु इति ललित कुमार त्रिपाठी वर्याः सम्प्रार्थ्यन्ते। इदानीम् अग्रिमसत्रस्य कालः सन्निकटः वर्तते, अतः अतीव संक्षेपेण अहं किमपि ब्रूवे। सर्वेभ्यः अत्र तत्र च विराजमानेभ्यः मम नमांसि। अत्र बहवः विषयाः आगताः, तेषु केचन बिन्दवः मया उच्यन्ते। प्रसङ्गतः अत्र हलन्त्यम् इत्यत्र अन्योन्याश्रये विचारः आगतः। तत्र केवलं सूचनामात्रा दिङ्मात्रं मया सूच्यते। पाणिनिना हलन्त्यम् इति सूत्रं यदा लिखितं तदा हल् इति पदं पारिभाषिकम् इति मत्वा कृतं चेदेव अन्योन्याश्रयः। किम् इदं प्रथमतया पाणिनिना एव प्रत्याहारः प्रयुक्तः? अत्र विचारणीयं सुधीभिः। वस्तुतः प्रत्याहाराणां विस्तारः अष्टाध्याय्यां पाणिनिना कृतः स्यात्, प्रत्याहार परंपरा तेन पूर्वतः प्राप्ता स्यात्। अच हल इति प्रत्याहारो कदाचित् पाणिनेः प्रागपि आस्तां, प्रसिद्धौ आस्ताम्। अतः पाणिनिना प्रत्याहार प्रयोगः अन्योन्याश्रयाय न कल्पते। रूढी तत्र अच इति हल इति पदस्य रूढी मंतव्या। अत्र अहं निष्प्रमाणं न वदामि। अत्र कश्चन आचार्यः मौनी श्रीकृष्णभट्टः सः नागेशात् परवर्ती वर्तते। तेन तर्कचन्द्रिकायाम् अयं प्रस्तावः प्रदत्तः यद् हल् इति प्रत्याहारः पूर्वं प्रसिद्धः प्रत्याहारः, अच् इति प्रत्याहारः पाणिनेः प्राक् वर्ती प्रत्याहारः, अनन्तरं पाणिनिना प्रत्याहाराणां विस्तारः कृतः स्यात्। केवलं प्रासङ्गिकं किञ्चित् अहं वदामि, अन्यत् किमपि। अनन्तरं आचार्यैः शुक्लमहोदयैः यदुक्तम्, अत्र विषयः वर्तते पाणिनियन् ग्रामर् एंड इट्स एप्लिकेशन्स। तैः एकं सूत्रमित्युक्ते बहु महत्वपूर्णः मन्त्रः शास्त्रकृतां यद्वचनरूपः वर्तते तदुक्तं यद् उच्चारणगौरवम् अपि च प्रतिपत्तिगौरवम्। अत्र किं गौरवं भवति अधिकं? वस्तुतः अत्र मध्ये मार्गम् अनुसरणीयम्। यत्र अतीव उच्चारणे लाघवम् आद्रियते, किंच प्रतिपत्तौ तस्य व्याख्यानार्थं पुनः दशग्रन्थाः अपेक्षिताः सन्ति चेत् तादृशः संक्षेपोऽपि नापेक्षितः। अपि च वक्तव्यं तु एकं वर्तते, तस्य निष्कर्षस्तु एकः बिन्दुः भवति। तदर्थं 10 घण्टानिमेषपर्यन्तं वचनमपि नापेक्षितम्। अतः अप्लिकेशन् तेषां वचनेन वस्तुतः अतीव महत्वपूर्णः पन्थाः तैः दर्शितः, येन सुगमपथा बोधः भवेत्, तावन्ति वचनानि वक्तव्यानि, अपि च अर्थगाम्भीर्यमपि भवतु इति अस्माकं कृते अप्लिकेशन् पक्षः। प्रत्याख्यानप्रसङ्गे तैः उक्तं प्रतिपत्तिगौरवविषये उच्चारणगौरवविषये अस्माभिः सर्वत्र आदरणीयम्। एवमेव प्रोफेसर भारतभूषण त्रिपाठिना यत् अत्र विभक्त्यर्थविचारे उक्तं यद्
आधारादिषु या कर्म संज्ञा क्रियते आधारादीनाम् अतिशिंस्थासां कर्म इत्यादिषु तत्र प्रयोगाः तथा भवन्ति अतः क्रियते। किञ्च अत्र विचारणीयम् अहम् आचार्याणां विनीत चैतन्य महोदयानाम् अत्र अभिप्रायं प्रकटयामि। मम अत्र स्वोपज्ञः विचारः अयं नास्ति यत् ते वदन्ति तत्र कश्चन अभिप्रायविशेषः निगूढः स्यात्। भवन्तः वैयाकरणाः विचारयन्तु। तेषामेव अहं वचांसि अत्र। उदाहरणं किं वर्तते? हरिः वैकुण्ठम् अधिशेते। अधिशेते इत्यत्र वस्तुतः हरिः वैकुण्ठम् अधिशेते। तत्र कदाचित् अधि इति अधिकारक्रियाम् अधिकृत्य शेते इति काञ्चित् क्रियां पूर्वं मनसि निधाय प्रयोगः आसीद् वा अनन्तरं सः अर्थः लुप्तः, प्रयोगः शिष्टः, प्रयोगः अवशिष्टः, अधिकृत्य इति अर्थः प्रयोगात् गतः, किञ्च प्रयोगस्तु आगतः। अतः अधिकारं विनापि प्रयोगः भवति। अतः कः मार्गः? कथाचित् अयं पन्थः एतादृशाः पन्थानः भवितुम् अर्हन्ति यत् पूर्वं प्रयोगः अस्मिन् अर्थे आसीत्, प्रयोगः इदानीं स एव वर्तते, अर्थः तादृशः नास्ति। तर्हि कः मार्गः? तर्हि पाणिनेः प्राक् अथवा पाणिनिकाले कदाचित् एतादृशः प्रयोगः आसीद् वा? एतादृशं सर्वत्र अस्माभिः अनुसन्धेयम्। एतत् सर्वम् अप्लिकेशन् दृष्ट्या भाषान्तरेपि कदाचित् अस्माभिः विचारयितुं शक्यम्। एवमेव तत्र आचार्यैः दत्तात्रेयमहोदयैः ये विचाराः अत्र उपस्थापिताः तेषु बहवः विचाराः वस्तुतः यथा एतैः उक्तं पाणिनीयस्य प्रभावः कुत्र? शास्त्रान्तरेषु पाणिनीयप्रभावः। वस्तुतः पाणिनीयप्रभावदृष्ट्या पश्यामश्चेत् तर्हि सम्पूर्णं पाणिनेः कालात् परम् अष्टाध्याय्याः परम् इदानीं ये केऽपि शाब्दबोध सिद्धान्ताः मीमांसकैः अथवा नैयायिकैः स्तुताः तत्र अर्धः अंशः पाणिनीयः एव वर्तते, अर्धः अंशः तैः कदाचित् कल्पितः। तत्र कारणं किम्? कारणमित्युक्ते तत्र पाणिनीयं शास्त्रं किं सर्वथा लोकम् अनुसरति? कदाचित् लाघवार्थं पाणिनीयं शास्त्रं लाघवं मनसि निधाय किमपि कल्पनामपि करोति। यथा इदानीं वयं संवृतप्रयत्नविषये पश्यामः। अकारस्य विवृतप्रयत्नविषये संवृतप्रयत्नविषये पश्यामश्चेत् तर्हि लाघवार्थम् इदानीं ह्रस्वः अकारः संवृतः अस्माकं स्वाभाविके उच्चारणे भवति। विवृतम् उच्चारयितुं शक्यः, विवृतरूपेणापि उच्चारयितुम् अ एवम् उच्चारयितुं शक्यः। एवमेव शास्त्रे अ इति उच्चारणीयः वा? किञ्च अस्माकं स्वाभाविकम् उच्चारणं भवति अ। तर्हि किञ्च स्वाभाविकं यदुच्चारणं संवृतम् उच्चारणं तदेव यदि स्वीक्रियते चेत् तर्हि पुनः प्रत्याहारदृष्ट्या या व्यवस्था कृता सा व्यवस्था न सिद्ध्यति। वस्तुतस्तु अकारोपि व्यवहारे क्वचित् शाखासु अकारः विवृतोपि उच्चार्यते, एवमपि उच्चारणं भवति। एवमेव ह्रस्वकारोपि भवति, ह्रस्व ओकारोपि भवति। किञ्च सामान्यमिदं व्याकरणं सर्वशाखाम् आश्रित्य तु न प्रवर्तते। सर्वासु शाखासु यत् सामान्यं तत् सामान्यं स्वीकृत्य प्रवर्तते। किञ्च संवृत विवृत विषये अकारे या व्यवस्था कृता यत् प्रक्रियावस्थायाम् एतद् पुनः तदर्थम् अ इति सूत्रं कल्पितं, पुनश्च पुरुत्रा सिद्धम् इत्यत्र सर्वापेक्षया तस्य सिद्धत्वं मतं तत् किञ्चित् शास्त्रीयम्। अतः पाणिनीयं यत् शास्त्रं तत् शास्त्रदृष्ट्या क्वचित् कल्पनामपि आश्रयति। अतः कदाचित् यत्र यत्र अनुभवाधीनं तत्र कदाचित् अन्येषामपि स्वीकृतिः भवति। कदाचित् क्वचित् व्याकरणशास्त्रे अनुभवात् भिन्नमपि शास्त्रीयं पक्षम् आश्रित्य किमपि कल्प्यते चेत् तत्र कदाचित् भेदः भवति। अतः मन्ये पाणिनीयशास्त्रस्यापि अर्धः प्रभावस्तु सर्वत्र प्रायेण दृश्यते एव सूत्रार्थानां प्रसंगे।
क्वचित् अनुभवम् आश्रित्य तेषां भिन्नः पन्थापि भवति। तस्मिन् विषये अहम् अधिकम् इदानीं वक्तुं न उत्सहे, समयः अत्यल्पः। सर्वान् अहम् इदानीं एवं वदामि, समयः समाप्तः, अतः ममापि समयः इदानीं पूर्णतः गतः, पूर्णतां गतः इति आत्मानमपि सूचयामि। अपि च अत्र येपि आचार्याः सन्ति तान् सर्वान् अहं घनतावचोभिः अभिनन्दामि। अथ च पुरतः उपस्थिताः ये आचार्याः सर्वान् प्रणम्य सर्वान् च अभिनन्द्य विरमामि। धन्यवादाः। ललित कुमार त्रिपाठी वर्येभ्यः अपि धन्यवादाः। अस्य विषये एकं वचनं त्यक्तं वर्तते, मया तद् अवश्यं वक्तव्यं। धात्वन्तरविषये यथा तैः उक्तं यद् येऽपि धातवः तत्र आदेशरूपेण अत्र उक्ताः, तेषामपि पृथक् रूपेण धातुता प्रयोगः आसीत्, अन्ये प्रयोगाः लुप्ताः। किञ्च कदाचित् एवमपि सम्भवति, धातु इत्युक्ते सर्वत्र सर्वे प्रयोगाः भवन्ति इति न। अतः स्वतन्त्रसत्ता धातूनां कल्पयितुं शक्या, किञ्च सर्वे प्रयोगाः तत्र सर्वे प्रत्ययाः सर्वे लकाराः प्रयुज्यन्ते इत्यपि न। अतः सर्वलकाराणां कल्पनां विनापि स्वतन्त्रधातुता सम्भवति। एतावता तृतीयं विद्वद् अधिवेशनं समाप्तं। समुपस्थितेभ्यः सर्वेभ्यः प्राज्ञेभ्यः पुनरेकवारं कार्यक्रमपक्षतः कृतज्ञतावचनानि वितीर्यते। हरि ओम्। अग्रे उपविशन्तु सर्वे कृपया। अग्रिमसत्रं तु अतीव विशिष्टं वर्तते। मल्टीडिसिप्लिनरी रिसर्च् इत्युक्ते संस्कृतं सङ्गणकम् इति भवन्तः सर्वे चिन्तयन्ति, तत् तथैव अस्ति च। अत्र हरि ओम्, कृपया कृपया उपविशन्तु। हरि ओम्, कृपया उपविशन्तु। So next session we will be having a demo of Sanskrit computational tools. So an international seminar on Sanskrit computational linguistics was held in Bangalore in 1987 actually. So after that, many institutions are working on Sanskrit computational linguistics. Many institutions are developing tools on it. See, for example, it started in Tirupati, now IIT Hyderabad, many IITs and many universities, Sanskrit universities are also working on it. So now we will be having many, how many demos, Chaitanya? We have 8 demos. So 8 demos from different various institutions from India and abroad. So I'll be Chaitanya. No, Chaitanya will start this. Sarvebhyo Namamsi. So we have Dr. Amba Kulkarni with us, who will be chairing this session. Can you please pin? Yes. Please wait for a moment. So let us begin. I will begin by giving a brief introduction about Professor Amba Kulkarni. So Professor Amba Kulkarni is the professor at University of Hyderabad. We all very well know.
in Department of Sanskrit Studies. She has worked extensively on Panini's Ashtadhyayi from computational perspective. She specializes in developing machine translation systems, morphological analyzers for Indian languages. She has initiated several computational tools, developed various computational tools where the concepts from Indian traditional grammar and logic in solving problems of contemporary relevance are applied. She has been working on developing Anusaraka among different pairs of languages and is working on applying Panini's grammar to different languages in the world. She is currently working on developing a dependency parser for Sanskritam. Her Sanskrit computational tools website is called as Samsadhani. All of you can visit on the browser. Is used extensively by students and teachers in India and abroad. So now let us enter into the session. So the first tool demo session will be provided by Dr. Kyoko Amano, who has joined. I would like to give a brief introduction about Dr. Kyoko Amano. Yes. So I would like to inform that Professor Amba Kulkarni will be chairing this session. Yeah. So I would like to introduce now Dr. Kyoko Amano. She is a researcher and lecturer at Kyoto University, Japan. She obtained her doctorate in philosophy in Indo-European historical linguistics in Friedberg University. She has also worked as associate professor at the Institute for Research in Humanities, Hakubi Center, Kyoto University. She specialized in the study of Vedic rituals, culture, and linguistics. So along with her is Dr. Hiraoki Natsukawa, who is a professor at Osaka Seikei University at the Faculty of Data Sciences. He obtained his PhD in the Graduate School of Engineering, Kyoto University, and is currently working as program-specific assistant professor and senior lecturer at the Academic Center of Computing and Media Studies, Visualization Laboratory, Kyoto University. He works on research in visualization and visual analytics to support understanding of big data and multivariate data. So let us welcome Dr. Kyoko Amano for her tool demo. Please go ahead. Yeah. Thank you for the introduction. Do you hear me? Yes, Yes, ma'am. yes, We are able to hear you. Thank you. And thank you for inviting me to this conference. Do you see my slide? Yes. So I would like to introduce our tool of visualization of the relationship among Vedic texts. And this is abstract. Our project developed a digital tool to visualize the relationship among Vedic texts using a mantra co-occurrence as a clue. In the graphs, we can observe which part in the selected two texts shows a close relationship to each other that can facilitate the examination of the internal construction and the development process of the Vedic text. We will develop a discussion about the background of the formation of the Vedic text. A mantra, you know, the ritual formula recited in Vedic ritual, it may appear in only one text, or it may appear commonly in several texts. The fact that it appears in common among texts can be interpreted as that there is a relationship between these texts. For example, two texts which have only few co-occurred mantras
can be observed as having far relationship. In this way, the co-occurrence of mantras allows us to examine the relationship between the text. We developed visualization of relationship, so an index of almost all mantras that appear in the Vedic text, indicating the text where the text they appear can be used as a data to enable a quantitative analysis of the co-occurrence of the mantras. This is Bloomfield, a Vedic concordance with new material added in Franciscini that is available in electric data. In a project, we extracted 19 texts from this data, focusing on Sanhitas, Brahmanas, and Aranyakas, and constructed the SQLite database of about 150 pairs of relationships among these references, and developed a visualization system to explore the relationship among them. This visualization system is a web-based application that runs on a web browser in a general PC environment. So the URL is this, Ancient India Natska Lab JP. So I show you now. So do you see the visualization graphs? Yes. Yeah, okay. Yeah, a table of the reference, the table is displayed above. They are arranged in Vedic schools. So Rig Veda, Atharva Veda, Sama Veda, Yajur Veda, etc. And love chronological divisions. The period 1 old to 4, relatively so later text. And 2 references can be selected from this list, and so click. Now Rig Veda is selected, but click and other text, then Atharva Veda Shaunaka here. Or click, then another text, click, then you can choose another text. Now we see the relationship between the between the Atharva Veda Shaunaka and the Kataka Sanhita. So then this is Maitrani Sanhita and Rig Veda. ऑलिव्हर बरोबर तीच आहे का ऑथर ते बघायचंय. Sorry? Please continue, ma'am. Okay. Okay. And the graphs are relationship between these texts. And one difference is displayed on the vertical axis. So here Rig Veda, is the vertical axis. In the another text, Maitrani Sanhita is horizontal axis. And starting with from the beginning, Rig Veda 1:1 to going to the end, and here Maitrani Sanhita 1:1 to the end, the 4th book. The co-occurrence of mantras in 2 texts is indicated by dot, here dot. And in this graph, this is parallel coordinate plot. The left side is Rig Veda and right side is Maitrani Sanhita. And the co-occurrence of mantras are displayed in line. Yeah. And in each figure, the correspondence can be checked by mouse over, then along mouse over, then you can see the text phrase, Rig Veda 647, etc. Yeah, and the axis from the beginning to the end can be reflect the internal structure of the text. When the dot or lines of co-occurrence appear in concentrated places, for example, here or here, Maitrani Sanhita 4th book, then they can indicate a close relationship
between the text. And the correspondence can be displayed for the entire text now in the entire text, but you can choose a certain chapter. For example, here, chapter column, and sorry for Japanese, but here, red and blue, and the red is now Rig Veda. So Rig Veda, 10th book, then you can see, you can get the data for the Rig Veda 10th book, or now blue, Maitrani-san hita, for example, 3rd book. Then you can get the data for the selected chapters in the books. And you can also select a certain ritual. So for example, you can choose here in this column in ritual, you see the names of rituals. So Agni Adeya, Advara ritual, Agni Chayana, etc., Agni Hotra, etc. And when you choose the Agni Chayana, then you can observe the mantras, only the mantras of Agni Chayana. So this feature facilitates the consideration of difference according to ritual. Calculation parameter of the calculation of each text is a number of mantras contained in that. The here 4,120 is a population parameter, and the number of mantras used in each ritual are displayed in this column. For Agni, for Agni Adeya, there are 60 mantras. For Advara ritual, 99 mantras, etc. And the displayed graph can be exported as a PNG image using this button, get a parallel plot and get scatter plot. So you can get the PNG data. Yeah, this is very useful. And the right part of the tool, yeah, the map displays a rough geographical location of the text, which is intended to allow the users to correlate the geographical location with the relationship among the text. So since this is currently just a hypothesis and very rough, so further research is needed to be able to show precise geographical data. So this is Sumimase, Tatra, we have a question. Hello. Yeah. Can I ask a question? Hi, yeah. Yeah. So yes. you mentioned about 150 relationships, right? So Yes. may I know what kind of relationships you are looking at? The co-occurrence of the mantras. Co-occurrence, but what are these 150 different types? I mean the 150 pairs. Yeah, 150 because we pairs. Yes. 50 pairs. So we selected here 19 text. So you can get the I 150 pairs. I got it. And another Yes. question is, can you use this for chronology purpose, deciding the chronology of various texts? Can you decide? Can you use this information, or have you used this information to decide the chronology of Vedic texts? This is hypothesis, just a hypothesis. Okay. And if we examine details, then we can improve this hypothesis and also these geographical locations. This is the purpose of this examination. Okay. Yeah. Thank you. Thank you very much. Are there any other questions? Are there any other questions from the audience? Yeah, we have a question here.
Yes. So the question is, what does the thickness of those dots indicate? Hmm? There are dots on the the left-hand dots, side. these dots are of different diameters. So Yeah. what does this diameter indicate? Yes. Hmm. You have in the scatter plot various Scatter plot, dots. yes. Yeah, in Yes. the scatter plot, there are dots or circles Hmm. with various dimensions, right? Ah, Some of them one. are small, some of them are big in size. So what Mhm. is what does this size indicate? This is the question. So many mantras, many Okay. co-occurring, many co-occurred mantras, then the big dot. Huh? Yes. So Okay. practically it's the same to the many dots, Okay. but Okay. we also express with a big dot. Yeah. Yeah. Hmm. So more overlap, the size is bigger. If there is less overlap, then size is smaller. Yes. Right? Yeah. Thank you. Thank you. Hmm. Chaitanya, are there any other questions? No, ma'am. We can have the next presentation now. Yeah. Next So tool. Yeah. who is the next one? Thank you. Thank you. Thank you so much. Thank you. Dr. Thank you very Kyoko. much. Yeah. Arigato. Thank you, Kyoko Amenu. So now we will have Dr. Anil Kumar from University of Hyderabad presenting his. Yeah. Yeah, there is another question for Dr. Kyoko, if she's around. I think, yeah, she is there. Yeah. Yeah. So is the website, can we access this website? The question is this tool available online? Can the public access Yes, it? yes. Yes, yes. Yeah. Okay. Thank you. Thank you very much. Hmm. Yes. So next presentation. Hello, madam. Can we use this tool to interpret Mahabhashya topics? Because in Mahabhashyam, in so many sutras, irrelevant topics also Sri Bhashyakara touches. So to know what are the topics exactly he touched, like that. See, as far as I understand, the tool that is developed is for the Vedic and essentially manually they have chosen the various texts and then with programs they have tried to find out where are the overlaps. So similarly for Mahabhashya, if you want to do, you will have to include Mahabhashya in this along with other texts, and the technology of course can be used, I think, because it's just That's finding what I wanted to know. yeah, it should be possible. So if you are interested in that, then you can get in touch with the authors and see if you can use their tools for your set of texts. Okay. Thank you. Okay. Yeah. Okay, Thank you very so much. thank you. We'll move on to the next presentation. presentation. Yeah. So the tool topic is, the demo is on START, Sanskrit Texts Annotation and Research Tool. Dr. Anil Kumar. Thank you, Chaitanya. Please allow me to share the screen.
Namaste everyone. I'm going to demonstrate Sanskrit text annotation and research tool. So in short, you can call it START. Um, it is a computational tool which is being developed by the Department of Sanskrit Studies, University of Hyderabad. Actually, if we see 10 years back, we started worked on e-readers, Sanskrit e-readers. So if you are familiar with the Samsadhini website, you can visit it and you can see. So here, Sankshepa Ramayana, Srimad Bhagavad Gita, Shishupalvadha. So like that, some e-readers are available. So this way you can see the e-readers. When we started work on it, we were doing it completely manually. So everything, each and every part we were developing manually. This shloka and this analysis, we have done manually. Now we are going to step up further. So now we have developed a tool, which is, its name is START. Using this tool, you can develop this e-reader automatically. Now, and what is and how it is working and how what is the history of this tool. So let me just brief it and I'll go to the demo part. So START provides a suitable user interface for the development of automated text semi-automatically needed for building e-readers. The backend of this START consists of an integrated Sanskrit computational linguistic platform like Samsadhini and the Sanskrit heritage platforms. Given a Sanskrit verse or Sanskrit sentence, START provides its complete analysis starting from the segmentation, morph analysis both way, inflectional and derivational, linking the nominal and verbal stems to various monolingual and bilingual dictionaries. And finally, the sentential analysis providing the Shabda Buddha pictorially. Means whatever analysis of the sentence is there, you can see it in a picture, in an image form, in a chart form. So that facility is also START is providing you. The user interface of START is also allows the user to edit the annotation. So whatever input or output you are getting through this tool, you can edit it. So the complete control of the data, editing, deleting, etc. will be in your hands. So that way you can use this tool. The edited annotation for a given text can be compiled automatically into an e-reader. So whatever data entry you are doing using START tool, you can see the result in Anusaraka format. So how we can do that? So let us start. You have to visit this home page of this START. So this is the URL. It is currently available online. You can also use it. But unfortunately, it doesn't work on mobiles at present. It works only on laptops and desktops. So to visit this website, you have to type this URL. And here we have given a guest login. You have to click on it. After clicking on it, yes. In future, yes. In future, yeah, you can use it on mobiles also. So after clicking on the guest login, you will take to the data entry form. So in data entry form, you will see that you will see on your left hand some input and output specific options. So at the beginning, you can see input encoding, means whatever input you are going to give to the machine. So that it's encoding you have to tell to the machine. So currently you can use Devanagari, Kyoto, Harvard, and IAST. So we are familiar with the Devanagari, so I'm using Devanagari. Similar way for output encoding also, you have to select the encoding. Then you have to go to the select source part. When you will click here, you can see test your own examples. That means you can give your own example also to the machine. And already we have given some sources to our machine, like Bhagavad Gita, Meghadoot, and Sankshepa Ramayana. So one of them you can choose. So I'm going to show you an example from Bhagavad Gita. Then after that, you have to select the chapter and then shloka number. Same problem he has. I think there might be some technical issue. Okay, let us take this one. Bhagavad Gita. Yeah. So when you will select the shloka number, automatically the particular shloka, the concerned shloka will appear here. Adhuna kinkaranam adhum adamim.
भवन्तः पश्यन्तु यदि धर्मक्षेत्र नाम कुरुक्षेत्र इत्यादि नाम एतस्मिन् श्लोके यदि किमपि सन्धिड् नाम सन्धियुक्तं पदमस्ति चेत् तर्हि आटोमेटिकली तस्य सन्धिविच्छेदोऽपि भवतु इति यदि इष्यते चेत् तर्हि तत्र सिग्मेण्टर् इत्यत्र आगत्य हेरिटेज सिग्मेण्टर् इति स्प्लिटर् इति स्वीकर्तुं शक्यते. Can you please zoom in? No, I'm Okay, fine. No issues. Yeah. No problem. and yeah, so suppose if you want to split your input, automatically you have to select to the heritage splitter, and after that you can go for the text type. So at present we don't have, but currently we are using this one. And then you can go for the text type. Text type means what kind of your input is. Is it Gadya or Padya? So that you have to mention. So if it is Shloka, then you can select the Shloka one. And then you can click on the show analysis. So you have seen, you just saw that after clicking, immediately it has brought the analysis. It is bringing because we have already saved into our database. So from there it is showing you. But suppose if it is not there in our database, then what to do? So for that, it will go to the Samsadhani website directly. I can show you also that. So let us first let us try to understand this example. After clicking show analysis, it will bring all the analysis. सर्वेषामपि पदानां पदविश्लेषणम् एतद् एवं रूपेण आनयति अत्र दर्शयति अत्र किं भवति इंडेक्स मध्ये तस्य पदस्य नंबर भवति नाम अत्र नंबर 1 अस्ति धर्मक्षेत्रे अत्र पश्यन्तु धर्मक्षेत्रे अत्र समस्तपदमस्ति परन्तु मशीन् द्वारा यन्त्रेण किं कृतम् एतस्य ऑटोमेटिकली तस्य तत्र मध्ये हाइफन स्थापितं यतोहि एतत् समस्तपदमस्ति इति ज्ञातम् अनन्तरं धर्मक्षेत्र सन्धिड् अस्ति तत्र मॉर्फोलॉजिकल अर्थात पदविश्लेषणं यत् अस्माकं टूल अस्ति तेन नानाविध तस्य विश्लेषणानि प्राप्तानि तस्मात् कांटेक्स्ट मध्ये तस्य तत्र किं विश्लेषणं भवति तदत्र आनयति ऑटोमेटिकली अनन्तरं तस्य एकं कारक रिलेशन नाम तस्य कारकं किं तदपि मशीन् कथयति अत्र एकः विषयः वक्तव्यः अत्र दोषोऽपि भवितुमर्हति तस्य दोषस्य परिहारः भवन्तः कर्तुं अत्रैव कर्तुं शक्नुवन्ति अत्र क्लिक् कुर्वन्तु नाम चिन्तयन्तु यदि धर्मक्षेत्रे अधिकरणं नास्ति विशेषणं नास्ति अधिकरणम् अस्ति तर्हि अत्र अधिकरणं टङ्कयितुं शक्यते So that is what I'm telling, sir. If it is wrong, you can edit it. Actually, what machine is doing, machine tries to identify relations automatically. Sometimes it may go wrong also. So that is happening. Actually, if I'll show one thing, I'll show the parser. Parser means Karak Vishleshan in pictorial way. So here you can understand. So I think it's a Visheshana of Kurukshetra. So that is why it is telling it's a Visheshana. So that is why it is bringing Visheshana. No, they're in generating level. Okay. It is विद्वांसः भवादृशाः विद्वांसः यदि एतेषां साधनानाम् उपयोगं कुर्वन्ति तत्र परिष्कारादिकं कुर्वन्ति तत् किं भवति तत् मशीन् अपि पठति तत् पुनः एतादृशं दोषं न करोति तत् अतः तत् सत्यमेव तदेव कथयामि no तत् पश्यन्तु no we are not feeding that's Please so here nothing is fitted machine is identifying automatically everything that is why I told you sometimes it may bring a wrong answer also so that you can edit it anyhow you can correct it it's the control of editing will be on your hand so that's not a problem for us but what machine is doing machine is trying to help you machine is helping this is not final final product no यन्त्रं सर्वमपि सम्यक्तया ददाति इत्येव नास्ति एतत् किञ्चित् साहाय्यमेव करोति यतोहि किमर्थं वदामि इत्युक्ते
अस्माकम् अत्र ध्येयः कः वर्तते, ई रीडर्स् निर्मातव्यम्, ऑटोमेटिकली ई रीडर्स् निर्मातव्यम्। तदर्थम् अत्र डेटा एंट्री किमपि करणीयं किल, डेटा एंट्री साक्षात् संपूर्णं हस्तेन मा भवतु, किञ्चित् मशीन् द्वारा स्वीकरोतु, तस्य प्रूफ् रीडिंग कुर्वन्तु, अग्रे गच्छन्तु, तथा अस्ति तत्र। अधुना मशीन् यत् किमपि आनयति तस्य सर्वमपि सम्यक् अस्ति चेत् सेव् कुर्वन्तु, अनन्तरम् एतस्य अनुसारक फॉर्मेट् मध्ये यदि रूपेण द्रष्टव्यं चेत् अनुसारक इत्यत्र क्लिक् कुर्वन्तु। अत्र पुनः पश्यन्तु, चैप्टर्स् आनीतं, नाम all the chapters are appearing. Now you have to click on your required shloka number and chapter number. So I did the data entry for this shloka. Just click on it. Now you can see it has converted all the data into Anusaraka format. So here you can see the colors. So each color means each color is assigned to one vibhakti. And here again you can show the parser, the karak relation here. And it can be also seen into various scripts also. Suppose if you want to see the complete data, complete e-reader into Telugu script, you just have to click on the Telugu script, do OK. Again you click on chapter 1, it will start to work in Telugu script. But the language will be in Samskrita. See. एवं रूपेण एतस्य सहायं स्वीकर्तुं शक्नुवन्ति। नाम एतत् किमर्थम् इत्युक्ते पूर्वं तु अस्माभिः ई-रीडर्स् इत्यादिकं सर्वं मैन्युअली कृतम्। अधुना एतत् सेमी ऑटोमेटिकली वर्तते। सेमी ऑटोमेटिकली इत्युक्ते किञ्चित् डेटा एंट्री क्रियतां, तस्य यदि किमपि प्रूफ् रीडिंग इत्यादिकं करणीयं चेत् तत् कृत्वा तत् सेव् क्रियताम्, अनन्तरं तस्य अनुसारक फॉर्मेट् मध्ये प्राप्यताम्। एतेन किं भवति, भवतां छात्राणां कृते तत् कार्यं दातुं शक्नुवन्ति। तम् एकं ग्रन्थं स्वीकरोतु, तस्य तत्र एवं रूपेण डेटा एंट्री कृत्वा एकम् ई-रीडर् निर्मातु। तेन किं भवति, ये एतस्य विषये अधिकं ज्ञातुम् इच्छन्ति तेषां कृते तत् साहाय्यं करोति। एतावदेव, धन्यवादः। तदुपरि अस्माभिः कार्यं क्रियते, अधुना एतावता न योजितम् इति। Have not fitted anything. It is bringing machine automatically. We are not doing anything. No database is there. It's working on Paninian grammatical framework. At present, we are giving the karak relations to you. So using these karak relations, you can go for the Shabdabodha. Because for Shabdabodha, you need karak relations, isn't it? So using these karak relations means like you can see the picture here. Yeah, this one. So using this pictorial image, you can go for the Shabdabodha further. We have not started work on that, but sure, in future we will work on it. Okay. अस्तु धन्यवादाः। Thank you very much, Dr. Anil Kumar. Yeah. So the next one. I think there are any questions? Yeah. Okay. Madam, question is this, that we are Indian, we are not going to tell for foreigners. Why always our scholars, those who are belonging from traditionally Sanskrit, they are telling Rig Veda, Yajur Veda, Sisupal Badha. So I don't know, I wanted to know it, that why we cannot say Rig Veda, why we cannot say that? To the question, this tool. If you have any questions related to the tool, please ask. Please ask any questions if they are related to the tool. Yeah, thank you. Yeah, okay. Yeah, asked. Okay.
Yeah, no, we agree. No, we do agree that correct pronunciation is necessary. Yeah. Yeah. Okay. Thank you. So let us move on to the next presenter, next demo session. It will be presented by Shri Jeevnesh Sandhan from IIT Kanpur. He is a PhD scholar. He'll be presenting on Samskrita Shala. PhD Jeevnesh Mahoday. You can start. There is a switch. So there is a question that you are doing PhD in which subject? So basically, I am from computer science background. So I'm doing PhD in CSE, Sanskrit Computational Linguistics. So we are developing tools, machine learning tools for the Sanskrit. I am working on developing tool models for the syntactic analysis, like segmentation, morphological analysis. Then we are also working on developing Anvaya system, which can do automatically. So all the models that we're working, they are on Anvaya, linear relation problem. So given the poetry, we will be getting the prose for that. So let me share my screen. I hope my screen is visible to everyone. Yes, yes. So today I will be presenting Sanskrit Shala tool. It is the web-based toolkit powered by deep learning for Sanskrit. I am working under the guidance of Professor Lakshmidhar Behra and Dr. Pawan Goyal from IIT Kharagpur. So why Sanskrit? Sanskrit is cultural heritage of India. It has got around 30 million manuscript and laudable efforts has been put for digitalization. But we find that it's limited usability due to lack of users language expertise. So many Sanskrit enthusiasts, those who want to understand the beauty of Sanskrit, but they do not have the strong background the way you people you are having. So how can we help them to get the understanding of that Sanskrit text? So for example, given any shloka, so how can we tokenize that? Then they compounding is ubiquitous in Sanskrit. So what are the semantic types of those compounds? Because that will eventually be needed to get the better machine translation. Then what are the dependency relation between the words they are present in the shloka? So in this sense, we need proficiency in a Sanskrit grammar. But many Sanskrit enthusiasts like me, they don't have such a strong background from Sanskrit. So how can we help them? For example, this is the shloka from Srimad Bhagavatam, Atma Ramasya Muniyo. So Chaitanya Mahaprabhu from the Gaudiya Vaishnava Parampara, he has given 61 interpretation to this shloka. So right, so can machine give at least some possible interpretation? So in this line, already some works already is going on. For example, the Sanskrit Heritage Reader by Professor Gerard Heard. So this toolkit helps to get the, this is the lexical driven toolkit and a rule-based system. So here, given any shloka, we can get its possible segmented solution and also the possible morphological analysis. There is another toolkit by Professor Amba Kulkarni, Sansadhani. So last session, so Dr. Anil was mentioning about this. So in this the same line, we are presenting this toolkit called Sanskrit Shala. So we ask this question that how can we utilize deep learning to provide ease making Sanskrit text more accessible? So currently we have developed a tool for the segmentation, morphological analysis, dependency parsing, and compound type identification. So I will just briefly
talk about what is the artificial intelligence that we are giving to these models. It will be very brief. If you need more details, so you can look to our papers that are already published. So this is the architecture of the model. It is the character level prediction. Given the input, so it will be predicting character level output. And you can see that here, the left hand side, these are possible solutions extracted from the heritage reader. And that solutions will be feeding to our model to get the correct segmentation for the given input. This is the another our model. This is for the morphological parsing. So here, this is the multitasking model. We are doing two tasks together, lemma prediction and also the morphological analysis. So given any shloka, raw text as an input, system will be able to provide its possible analysis. And recently, hackathon was organized by University of Hyderabad, and there this model stood first in the leaderboard. And there is another model, dependency parsing model. So this model also currently reports the state-of-the-art results. So we have some training data, development set data, and test data. On that test data, so we train on training data, and then we evaluate and test data. So there are multiple approaches proposed in the literature, and compared to that, our proposed approach is reporting the best result. And finally, this is our model on the compound type identification. So this compounding is the context sensitive phenomena. For example, aham pitambaram namhami. So pitambaram, there are two possible semantic roles, like Tatpurusha also possible and Bahuvri also possible. So it depends on the context, in which context that particular compound is used. So we have developed the model which is context sensitive. So it will also consider context and it will try to give the solution. But one announcement that all these models that we have developed, they are not 100% correct. Whatever the training data we are getting, based on that we are developing and trying to improve. So eventually, this is the initial start, and eventually we will be having the more powerful models, which will do most of the, which will give most of the solutions correct. So this is our toolkit. So I will just try to show you. I hope you'll be able to see my screen. Okay, great. So this is the toolkit. This is publicly available for access. You can also try it and work it out. I will share the link in our WhatsApp group. Just have a look. So for this toolkit, we are also giving the rule-based chatbot. At left side, you can see that it will make you familiar about this tool, like how you can use it. Some simple frequently asked questions are feeded here. This is the rule-based system. You can find like solutions. What is this? What are the possible uses of these, and like that. So that answers you can get from here. And here you can see that all these four models, they are here integrated, and you can just go and click on it, and you will get such a window where you can give input to the system. So let us try with this example. So, so what we'll do now, given this input, system has gone to the heritage reader. These are the possible solutions. These are the possible solutions given by the heritage reader. So now, but heritage reader not telling what is the exact correct segmentation. So our model, which is trained using the data, so it will show what all possible, what are the correct solution as per him, as per the model. So that correct solutions are getting highlighted here by yellow. You can see yellow blinking. So here there are multiple same words are there because due to morphology, like there are some segments of compounds and some are individual words. So let us select the words which is our system is suggesting as a correct. So this is the final segmentation, and you can see if you want, you can also download it. So this is about the segmentation model. Let me go to the another model, which is morphological analysis. Please conclude in another 4 minutes. Okay, sure, fine. So similarly, okay, fine. So similarly, this is the module for the
morphological analysis, there is model for the dependency parsing. The given a shloka system will predict. And in case there are some mistakes our machine is doing, so we can remove those tags and add the new tags, whatever possible. So that facility is also there. And once you correct that, you can store it, and then same data can be used to retrain the model to make them more powerful. And similarly, we have this segmentation, sorry, the compound type identifier, which will be context sensitive. So before concluding, let me have the final slide here. So currently we are working on the analysis of the composition by Chaitanya Mahaprabhu. Its name is the Shikshastakam. So we are, because this Shikshastakam is the a backbone of Gautya Vaishnava Sampradaya, like they are the main teachings of this Sampradaya. And Chaitanya Mahaprabhu was known for his expertise in Sanskrit. Also, I have shown you the one shloka, Atma Ramasya Munyo. For that shloka, he has given the 61 possible interpretation, and there are so many such miracles he has shown for his Sanskrit expertise. So this is the only composition that is available till now. So only it is 8 shlokas there available, and we are interested to explore the hidden beauty of this composition. So for that, we are looking into different aspects like metrical analysis, alankar analysis, and dhvani, like how deep meanings are there. So for that, we are looking for experts, those who can help from this poetry, domain, literature. If you know, if some of you are here who can help us to give input for this, or if you know some colleagues, so please connect them to us. This is my contact and also contact address. If you want to personally talk, so I am here. So this is all about our tool. So if you have some questions, clarifications, so you are feel free to ask. Yeah. That was wonderful presentation. Thank you very much. Do we have any questions here? Yeah, please go ahead. How do you see the future of your tool to train Sanskrit beginners? Because the Sanskrit library, I represent that institute. We have developed a Shabda Brahman online exercise tool where the learner gets automatic feedback. You are showing here, I think prerequisite is somebody knows Sanskrit. Yeah, so currently we are targeting for the audience who have little some familiarity with Sanskrit, but not the experts, like very much expertise. So they are interested a little bit, and to help them, like to facilitate them the way, for example, Samsadhani or Heritage Reader, they are showing that these are the possible solutions and you can choose from them. So mostly the audience is those who are a little familiar with the Sanskrit for the initial phase. And eventually, once the model gets powerful enough, then we can release them for everyone. Okay, thank you. We have one more question there at the back. So currently in the back end, which particular programming languages you are using, and what is the precise reason for that, and why not others? So can you please briefly explain about? All our models, they are built using the Python framework. So Python is very much used these days for deep learning, and all the available toolkits like the TensorFlow and PyTorch, all they are developed using this language. That's why we have preferred building on Python. Thank you. So shall we move to the next one? Yeah, thank you. The next tool demo will be presented by Shri Ankit Mishra, who is a PhD scholar in Central Sanskrit University, Gangaraj Jha campus. Presenting please move to a silent location.
No, we are unable to hear you. Please move to a silent location. We will take your presentation later on. The next tool demo will be presented by Shri Sudhanva Manjunath and Shri Abhay Pratap Singh. Please introduce yourself and then you can proceed. सर्वेभ्यः नमो नमः। मम नाम सुधन्वः आत्रेयः। अहं संस्कृतेन वर्तुं न शक्नोमि इत्यर्थः आङ्ग्लभाषायां ब्रवीमि। Okay, it's nice to meet you all here. I'm Sudhanva Matreya and I'm a bachelor's student. I'm doing my third year in computer science in Reva University, Bangalore. Myself, Abhay. I'm also in same university, Reva University, Bangalore. We have developed a tool called Kailasa. Kailasa is basically a Sandhi Vibhajana website. It performs the Sandhi Viched once you have given the input and recognizes the Sandhi. And let me tell you the background of this work. Initially, one of our teachers asked us to work on one of the projects it's this project. You can see that this is the Kashmiri script known as Sharda. Sharda is currently a dead script. No one actually uses it. And most of Kashmiri is written in Arabic. And we wanted to revive this script. And for that, we needed some basis for the translation and all other Sanskrit grammar. So we started looking into Sanskrit grammar and we thought that we'll create a site based on Sandhi Viched. And that's when we came up with Kailasa. So I can read that Kailasaha Tantra Shasadanam Shabdam Vibhajya Sandhir Nama Likati. So it's basically the site which performs the Sandhi Vibhajana and gives you the Sandhi name. So you can see the pipeline over here. We are using a Streamlit UI, and then we are actually converting the text to the text input is in IAST. IAST is the International Alphabet of Sanskrit Transliteration. So currently we are using a state-of-the-art model by Oliver Helwig. As we couldn't use our own unsupervised learning model, it's under work.
So like we are using Oliver Helwig's state-of-the-art model. So like it basically takes text in IAST form. So we convert the IAST text to Devanagari and Devanagari text to IAST so that we can get the exact Shabda. Okay, you can see that like once we give the text, it gets converted to Devanagari and then it's sent to the Sandhi split model. And then the Devanagari is converted to IST back and then it's sent to the vowel recognition part where we recognize the vowel. Yeah, so like we are currently using this table since we are not very proficient with Sanskritam. So we went like, if the first letter is A and the second one is also A, we're going to get like Savarna Dirgha Sandhi. So that's the logic that we are using as of now. Can you please show the tool, actual tool? Yeah, I'll show it once the presentation's done. Yeah, no, because totally we have 10 minutes. That's Yeah, yeah. I can manage it. Yeah. So like once the vowel recognition is performed, we send it to the Sandhi recognition module where the Sandhi recognition takes place. So like a little more about the model that we are using. We are using Oliver Helwig's model. We can see it here. You can access the model over here. And like also we are currently targeting for Swara Sandhi. And we also compared with the existing tools. Like one of the tools is JNU tools and another one is University of Hyderabad Sandhi tools. And we achieved a higher accuracy compared to those. We got like 70 to 80% accuracy when splitting the Swara Sandhi words. And then you can consider the key points to be noted. Like the IST to Devanagari conversion script is actually like O log n time complexity, which is better than the current tools, which gives you O of n time complexity. And then again about the Oliver Helwig model. And I'll just show you a demo of the tool. Okay, so that here you can see the UI, we have the contact page, FAQ section, and then like here are some examples which I wanted to show to you. So like the Devanagari text is converted to the IAST form. The background, you can see that it's converting everything and it outputs the Sandhi, like Pustakalaya is Pustaka Alaya, and then it gets converted to Devanagari in the fourth step. And then you have and the vowel recognition. And then in the last step, the Sandhi is being recognized. And if you want to like perform the Sandhi Vibhajana on multiple words, you can actually use this. And like the model, like the entire pipeline consumes around 7 seconds to perform the Sandhi Viched and the recognition. But the model is actually like, it takes around like 2 to 3 seconds to perform the entire procedure. You can see the IAST text over here. And then the Sandhi text over here. And you can see that most of the words are actually split properly, but then the model is like around 70% accurate as of now. You want to say anything about it? Any questions? We actually used the huge data set of IAST text words, and then we ran it. Like we ran it multiple times, and then we found the accuracy was around like 68 to 70%, which is better than the current Sandhi tools. And then the time complexity is also less, so it actually computes faster than the existing tools. Well, I have a set of questions and some clarifications also. You said that you have compared it with the University of Hyderabad Sandhi splitter. Actually, our Sandhi splitter is almost 15 years old. We have stopped working on it.
because already Professor Gerard Huet has developed much efficient Sandhi splitter. This is just a comment. Just that I wanted to say that the comparison that doesn't make any sense. The second point I would like to mention about is typically in Sanskrit, we come across multiple possibilities of splitting. So there is a slasha or ambiguity, and you can split a given word in several different ways. What I see from your tool is it produces only one analysis. So how will, is there any mechanism, or have you thought about handling or producing multiple answers as well? Actually, the corpus which is being used in this model has the multiple Viched Shabda too, but then like we are No, not not showing it in this multiple example. shabdas, multiple splits, Yeah, that's multiple what, like, ways of splits. you're trying to say that like there are 3 combined words, right? No, not 3. No, I'm not saying that. Same word XYZ can be split as X1, Y1, Z1, or X2, Y2, Z2, or X3, Y3, Z2, or maybe A, B, C, D, whatever. There are multiple possible ways of splitting. For example, Shveto Dhavati, Shveto Dhavati, Shva Itah Dhavati, or Shvetah Dhavati. These are 2 different ways of splitting. So do you have this mechanism of producing multiple possible splits? Like I mentioned in the beginning, like we are still working on that unsupervised model, and currently we are performing dictionary-based brute forcing. Okay. So like once we are done with the unsupervised model, it will be able to give you the multiple splitting. I don't know. Well, okay, fine. Okay, thank you very much. Any other questions? Yeah, one more question. So is this tool open source so that others can do performance testing or something? Yeah, it's published on GitHub. I'll share the link. Fine, sure. Thank you. No, actually, like I said, the accuracy is 70%. So I didn't want to give a wrong word over here, which doesn't perform the splitting. So I just have a list of words which is working accurately. Okay, thank you. Yeah, only on the 70% of the words. Okay, yeah, thank you. Thank you very much. Now we'll have the next thing. Shri Ankit Mishra has joined again. He's ready. Okay. Let us have Shri Ankit Mishra, who is a PhD scholar from Central Sanskrit University. Can you please try again? Ankit Mahoday. If you have joined from 2 devices, please join using only 1 device. हरि ओम सम्प्रति ध्वनिः आगच्छति इदानीं समीचीनमस्ति कथयतु क्षम्यतां किञ्चित् असुविधा जाता अतः अस्तु येऽपि सन्ति सभागारे विद्वांसः समुपस्थिताः तेषां चरणयोर्मध्ये सततं प्रणमाम्यहम् सततं प्रणमाम्यहम् भारते मे भवद्जन्म संज्ञाङ्कितजनाः ननु परिसरस्य शोधार्थी आशीर्वादं ददातु मे आशीर्वादं ददातु मे। ये मैं माहेश्वर सूत्र पर अपना जो है कुछ प्रोग्राम लिखा हूँ। ये एक प्रकार से टूल पूरी तरह से नहीं है। इसमें हम संस्कृत, मैं पूरा संस्कृत फील्ड से हूँ, पूरी मेरी पढ़ाई परंपरागत हुई है, तो हम संस्कृत छात्रों को
प्रोग्रामिंग में बहुत समस्या जाती है। जैसे कल आदरणीय गुरुजी ललित गुरुजी चर्चा कर रहे थे कि हमको यदि एमए में ही कुछ प्रोग्रामिंग के विषय में, कुछ गणित के विषय में यदि सिलेबस के माध्यम से यदि हमको पढ़ाया जाए तो आगे इस क्षेत्र में हमको इतनी समस्या नहीं जाएगी। तो इसी दिशा में आदरणीय ऋषिकल्प चैतन्य सर ने कहा कि संस्कृत छात्रों को कितने सरल तरीके से प्रोग्रामिंग सिखाया जाता है, तुम इस दिशा में काम करो। तो अभी रुचिकर तरीके से मैंने माहेश्वर सूत्र को लिया है। आप उसमें कोई भी प्रत्याहार का नाम डालेंगे तो वह इत संज्ञा होकर के उसका लोप होकर के आपके सामने आउटपुट में प्रत्याहार आ जाएगा। और माहेश्वर सूत्र के विषय में पाश्चात्य विद्वानों ने बहुत विचार किया है, जैसे कि आदरणीय किपारस्की जी, इन्होंने जो है रसायन शास्त्र पर आधारित ये कैसा हो सकता है, इस दिशा में माहेश्वर सूत्र पर काम किया है। किपारस्की जी, क्षमा चाहूंगा, मेंडेलवी जी, इन्होंने केमिस्ट्री को लेकर के, और किपारस्की जी इकोनॉमी एंड द कंस्टिट्यूशन ऑफ द शिव सूत्रास, इस विषय को लेकर के माहेश्वर सूत्रों पर काम किया है। और से बहुत वेब के पीटरसन जी गणित पर लेकर के इन्होंने काम किया है। अर्थात बहुत पाश्चात्य विद्वान माहेश्वर सूत्र पर काम किए हैं और अपने भारतीय विद्वान तो काम किए ही हैं। तो हम माहेश्वर सूत्र को अभी देखेंगे। तो मैंने यह जो प्रोग्राम किया है, तो एक तो आप सीधा आउटपुट देंगे, इनपुट देंगे तो वह आउटपुट आएगा टर्मिनल के माध्यम से। तो मैं आपको यह अपनी स्क्रीन शेयर करके दिखाता हूं। ये जैसे मैंने टर्मिनल ओपन किया, आई होप ये मेरी स्क्रीन शेयर होने लगी होगी। रही है। जी जी, थैंक ओके। थोड़ा सा मिस्टेक कर दिया मीनिंग में, क्यों आई। अंकित, आपका जी, शेयर नहीं हो रहा है। वो अभी बोले कि शेयर हो रहा है। नहीं, मुझे दिख नहीं रहा है। थोड़ा स्लो है, स्लो लोडिंग अच्छा, ऐसे दिखा स्लो है, रहा है। ठीक हाँ, जी। ठीक है। तो ये मैंने यहाँ पर आया, हाउ मेनी प्रत्याहार डू यू वांट, जी, मतलब अंकित आप जी, जो है। अंकित जी जी, हरिओम। आप एक बार हरिओम। स्टॉप शेयरिंग करके फिर से शेयर कीजिए। ओके ओके, थैंक यू। ये मैंने पुनः किया, अब दिखा रहा है। नहीं नहीं जी, नहीं नहीं दिख आ रहा। रहा है। डबल क्लिक करके देखिए। जी जी, नहीं, दिख नहीं रहा आपका स्क्रीन। अच्छा, स्क्रीन नहीं आ रहा। आप डेस्कटॉप शेयर करिए। एक मिनट, मैं कर रहा हूँ। हाँ, एक मिनट में मैं कर रहा हूँ, अलाउ करिए। अलाउ करिए। किस पे चले? ये टर्मिनल भी चलाना है। हाँ, दोबारा ज्वाइन, ये फायरफॉक्स क्रैश हो रहा है। कहाँ लिंक कहाँ?
महोदयः इदानीं कर्तुं शक्यते वा अन्यथा अनन्तरम् अपि स्वीकर्तुं शक्यते एतदनन्तरम् इतोपि एकम् अस्ति एकं वा द्वौ वा अस्तु अग्रे स्वीकुर्मः अग्रे अस्तु अनन्तरं करिष्यामः नहीं हट हटा अंकित, आपकी आवाज नहीं सुनाई दे रही है। आपको पूछा जा रहा है कि बाद में आप कर सकते हैं। वो शायद नेटवर्क की कुछ प्रॉब्लम होगी। आई थिंक वी शुड गो अहेड विद द नेक्स्ट वन एंड वी विल गिव हिम opportunity later again. Okay, yeah, so go ahead with the next one, Chaitanya. Yes ma'am, thank you. We'll move on to the next one. The next tool presentation is on Sanskrit spell checker. It is presented by Shri Prasanna Venkatesh, who is a PhD research scholar in the Department of Sanskrit, Ramakrishna Mission Vishwavidyalaya. Namaste, am I audible? Hello? Am I audible? Yes, yes, you are audible. Little sound should be little more. Increase the volume. Is it okay now, ma'am? No, no, it's very feeble. Probably you're on mute. No, it's no, ma'am. Yeah, now it is audible. Yeah, now it is okay. Yeah. Hello? Yes, yes, please go ahead. Hello, ma'am. Yes, yes, you are audible. Please go okay. ahead. Now is it audible, ma'am? Yes. Yes, okay. आगतेभ्यः विद्येभ्यः नमो नमः नमस्तदसे. So I'm doing my PhD. My name is Prasanna Venkatesh. I'm doing my PhD in the Department of Sanskrit, Ramakrishna Mission Vivekananda College, Chennai, under the guidance of Dr. S. Muthu and with the help of Dr. Amba Kulkarni. So as a part of my PhD, I'm working on a spell checker for Sanskrit. So why do we need a spell checker for Sanskrit? So with the current advanced language technologies for all other languages, people, users expect a spell checker, grammar checker for Sanskrit. So it is a fundamental tool for text editing and daily usage also. Other than that, editors who are there are a lot of books and magazines published in Sanskrit, so a spell checker would be useful for them too. And scholars who are writing new compositions, it will also help them. Then students, we have research students, research scholars who are writing their thesis and articles also in Sanskrit, so it will help them write without any mistakes. Then a spell checker can also be used for correcting OCR mistakes. After the text is we do OCR on the text, it can help in correct the mistakes there also. And a spell checker can also help new learners in Sanskrit to learn correct spellings of the word. So I'm using Hunspell for developing the spell checker, mainly because it is a popular spell checker, and it is integrated into many existing softwares that users already use. For example, Firefox, Mozilla,
Firefox, Google Chrome, LibreOffice. So when we have a spell checker for using Hunspell, we can have the Hunspell is tightly integrated into all these softwares. So when we develop a spell checker for Sanskrit using Hunspell, then people can enjoy the spell checking support in the platform itself. They don't have to go to an external website or external app to just for spell checking. So currently I'm using the Hunspell. I have developed a web interface. I'm going to demo the web interface now. The website is open, is for public use also. It can be accessed to using the URL displayed here. I will go to the spell checker, online spell checker. So in the screen, in the text box, this is the box. So in the text box, we have 4 sentences. So as we can see, there are no spelling mistakes in any of these 4 sentences. But what if we write a wrong sentence, a sentence with words which have spelling mistakes? For example, let me write So in all the 3 words here, we have spelling mistakes, which we commonly make because of the phonetic keyboard that we use. So for example, instead of writing Visarga, we may write H and it will come in it will result in Ha. So the spell checker correctly identifies, the interface correctly identifies that Ramaha is wrong. And when we click on the word, it offers suggestions to correct the mistake. So we have Ramaha in the first suggestion itself. So we click Ramaha, and when we click it, the word is replaced with the correct spelling. Similarly, Sita Yaha is wrong. There is no word Sita Yaha. So the possible words are Sitaha, Sita Yaha. A spell checker cannot know which is the correct word without knowing the context. Since a spell checker cannot know the context, it offers both the suggestions, Sitaha, Sitayaha. We can choose based on the context. Here, Sitayaha is correct, so I select Sitayaha. Similarly, Pathihi, instead of Ti, I by mistake typed Thi, so it resulted in Pathihi. So we can click on that and correct the word also. Similarly, if we might sometimes miss a few letters. For example, instead of Mamakaha, we may write Mamkaha because we forgot to click A by mistake. So even clicking on that, we have suggestions: Mamakaha, Mamikaha, etc. You can select Mamakaha. You can also correct word spelling mistakes, which are so the whatever we usually make mistakes using a phonetic keyboard or an inscript keyboard, or the spelling mistakes that occur in OCR. So those things are handled. Those things are also handled. So for example, there is a common mistake of writing Devena instead of Devena. So this is a common mistake, and so it will also mark that as an incorrect word, and we can use we can click on it and select the correct word. Similarly, Ramena instead of Ramena, that is also corrected by the spell checker. Using the spell checker, we can correct it. There is also another thing. As I said before, a spell checker can help beginners learn the correct spellings of words. For example, let us say Guruhu Sikshati. We know Sikshati is wrong because Sikshati is a Siksh Dhatu is an Atmanipati Dhatu, so it should be Sikshate.
But a new beginner in Sanskrit will not know that the correct form. So sometimes spell checker can a simple spell checker can help in correcting the grammatical mistakes as well as helping the users learn the correct usage of the word. Here in the suggestion we have sikshate as the correct word. So as we can see here, whenever we write anything, we have any spelling mistake in the text, it will correct and it will mark it with a red underline and show when we click on it, it will show the correct suggestions. Currently only the Kartari forms of all the nouns are supported, and most of the nouns from the dictionary are supported, and Kartari forms of the verb forms are supported. Currently compounds are not supported. Like if you have a very long compounded word, it will mark it as incorrect, but though it may be incorrect, but we will add support for it in the future. We are planning to add support for it in the future. Can you there are please conclude yes. in another 1 or 2 minutes? Yes, it's almost done. And for example, if we make a mistake here, aham gramam, we know this is wrong because of monuswara. Because of monuswara, it should be anuswara but not makara. But since it is dependent on the word which is following next, such errors cannot be identified by the spell checker. We need a more a grammar tool like that for identifying such spelling mistakes. But aham, the makara and the anuswara, both forms are valid, so it is a correct word. But it cannot identify mistakes based on the words coming next to it. So these are some limitations. That's it. So thank you for listening. I'll be happy if there are any questions. Thank you very much for presenting. Do we have any questions from the audience? Okay. Can we have remarks from the chair, ma'am? Yeah. Yeah. So any other presentation or all presentations are over? Namaste. Now Vidwan Chaitanya will present our computational tools website from Karnataka Sanskrit University, Sambhasha. I request him to take 2 minutes according to his own request. Thank you very much. Namaste to everyone present here and through online. I'll be presenting the screen. Able to see the screen? Okay, I think there is some delay. Yeah, this should be fine. Okay. So my name is Chaitanya Lakkondi. So I'm a PhD research scholar from Karnataka Sanskrit University, Bengaluru. We at KSU, Karnataka Sanskrit University, we are a team of computational linguistics researchers who have expertise from various fields, including traditional grammar, modern fields of engineering, and a mixture of both the fields. So our team comprises of people from all these various backgrounds.
अतः अत्र बहवः जनाः कार्यरताः सन्ति ये आधुनिकविद्यां पठितवन्तः पुनश्च पारम्परिकपद्धत्या व्याकरणम् अधीत्य आगतवन्तः तथापि जनाः सन्ति। अस्माकं गणः एवम् अस्ति। अस्माभिः बहूनि कार्याणि क्रियन्ते। अत्र केवलं मया दिग्दर्शनं क्रियते तावदेव समयस्य अभावात्। संभाषा इति अस्माकं गणस्य नाम। संभाषा अर्थात् संगणकभाषा। तत्र केनचित् विदुषा उक्तं संस्कारगुणसंयुक्ता सम्यग्ज्ञानप्रकाशिता अतिभाषा संभाषा इति उक्तमस्ति। अतः संभाषा इति अस्माकं गणः। अत्र संभाषा.ksu.ac.in इति लिङ्क् परिसन्धिः वर्तते, सङ्केतः, जालपुटस्य सङ्केतः वर्तते। अत्र होम् कोर्सेस् प्रोजेक्ट्स् इति बहवः तत्र प्रक्रमाः वर्तन्ते। Let us go to projects. I would like to briefly show 2 or 3 projects. The first one is the Vyakarana related project, that is Namadhatu Rupika and Namadhatu Nishpadika. The project essentially is to derive the Namadhatu Rupani, Tinganta Rupani, but formed using Namadhatus. So here we have Namadhatu Vishleshika and Namadhatu Nishpadika, 2 forms. Let us go to Namadhatu Nishpadika. Here we need to enter the Pratipadikam. Adau atra Pratipadikam deyam. Putra, Shala, Kavi, Rajan. Tra Pratyayaha aneke bhavanti. Kyach, Kamyach, Kyang, Kyash, Kvip, Ning, Nich ityadayah pratyayaha. Bhinna bhinna artheshu bhavanti. Samanyarthe, Utkatarthe evam bhavanti. अहं सामान्यार्थे क्यच् प्रत्ययः कथं भवति इति दर्शयामि। इच्छार्थे, सामान्य इच्छार्थे वि इति अस्ति प्रातिपदिकं, क्यच् प्रत्ययः सामान्य इच्छार्थे। सबमिट् इति कुर्मः। अत्र कवि प्रातिपदिकं प्रत्ययः कवीय इति नामधातुः आगच्छति। परस्मैपदं धातुः। तत्र कवीयति, कवीयतः, कवीयन्ति एवं प्रकारेण रूपाणि निष्पद्यन्ते। तथैव यदि कवीयामः इति रूपं दीयते चेत् तस्य विश्लेषणम् अपि आगच्छति। एवमस्ति प्रथमं। द्वितीयं तावत् भवति पाली टु संस्कृतं मशीन् ट्रान्स्लेशन् टूल्। तत् अत्र विदुषी स्वाति महोदया अत्र अस्ति। स्वाति महोदयया मशीन् ट्रान्स्लेशन् टूल् महोदयायाः PhD कृते कृतमस्ति। तत्र पाणिनियन् ग्रामर् अथवा पाणिनियं व्याकरणम् उपयुज्य तानि सूत्राणि अथवा नियमान् उपयुज्य कथं वा पाली टु संस्कृतं ट्रान्स्लेशन् कर्तुं शक्यते इत्यादि विषयेषु PhD आसीत्। तस्य टूल् अपि उपलभ्यते। तस्य एकम् उदाहरणं दर्शयामि झटिति। साङ्गणिकपाळि इति तस्य नाम। पाली कंप्यूटेशनल टूल्स। अत्र होम पेज अस्ति। तथागतो धम्मं भासति। अत्र सबमिट कुर्मः। तथागतः धर्मं भाषते एवं ट्रान्स्लेटेड आउटपुट आगच्छति। अत्र सामान्यः प्रश्नः अस्ति, सर्वेषां वाक्यानाम् एवं भवति वा इति प्रश्नः भवति। सत्यं, तत्र अस्माभिः फाइनाइट स्टेट ऑटोमेटा इति किञ्चित् प्रक्रमः, कश्चन प्रक्रमः उपयुज्यते। तत्र डेटाबेस मध्ये पदानां यदि मॉर्फोलॉजिकल एनालिसिस अस्ति, नाम तेषां व्याकरण अंशाः, नाम तस्य लिङ्गं प्रातिपदिकम् इत्यादिकं भवति चेत् डिक्शनरी वतेव, न तु सम्पूर्णं वाक्यं न भवेत्। तत्र डिक्शनरी मध्ये सम्पूर्णं वाक्यं स्वीकृत्य अस्माभिः ट्रान्स्लेशन् एतस्य वाक्यस्य अयम् अनुवादः एवं न भवति। तत्र व्याकरणस्य अंशाः तत्र स्वीकृत्य एव तत् ट्रान्स्लेशन् अनुवादः भवति। तस्य इतोपि विवरणं सर्वम् अपेक्षितं चेत् भवन्तः स्वाति महोदयां प्रष्टुमर्हन्ति। अस्तु, इतोपि एकं दर्शयामि। तत्र
अस्तु अन्वयचित्रणम् इति एकः तन्त्रांशः अत्र दृश्यताम्। किं भवति यथा पूर्वम् अपि दर्शितं तत्र अनिल महोदयेन दर्शितमासीत् कारक डिपेंडेंसी पार्सर इत्यादिकं दर्शितमासीत्। आम् तस्य मैनुअल रूपेण नाम अस्माभिः एव एतत् सर्वं कथं निर्मातव्यं चित्रम् इति अत्र टूल अस्ति। अत्र नोटेशन सर्वं तु डॉक्टर अम्बा कुलकर्णी महोदयायाः एव नोटेशन तत्र कार्यं परिश्रमः अस्ति। तत्र अस्माभिः तदेव स्वीकृतं यथावत् स्वीकृतमस्ति। वस्तुतः एवं प्रक्रमः ऑटोमेटिकली कर्तुं शक्यते। तत् अम्बा मैडम्स् महोदयायाः तत्र संसाधनी मध्ये उपलभ्यते। परन्तु अयं प्रक्रमः किमर्थं कृतः इत्युक्ते मैनुअली पृथक्तया नाम अत्र 1 to 7 अत्र पदानि विद्यन्ते। अग्रे सम्बन्धः विशेषणम् इति अस्ति। 6 इत्यस्य अर्थः षष्ठे पदे तस्य सम्बन्धः, विबुधः सखः इत्यस्य सम्बन्धः नृपः इत्यत्र अस्ति इति द्योतयति तत् नोटेशन चिह्नीकरणम् एवमस्ति। डायनामिक एव अस्ति। डायनामिक इत्यस्य ड्रा इति क्रियते चेत् रियल टाइम इदानीमेव आगच्छति। सामान्यवाक्यं रामः वनं मास्तु अयोध्यां गच्छति इति कुर्मः। रामः अयोध्यां गच्छति। अस्तु स्प्लिट वर्ड्स इति दीयते चेत् रामः अयोध्यां गच्छति। इदानीं रामः अस्य कर्ता भवति। कस्य? गच्छति इत्यस्य गमनव्यापारः। अयोध्यां कर्म इति स्वीकुर्मः। 2 3 ड्रा इति क्रियते चेत् इदानीं रामः अयोध्यां गच्छति। कर्तृत्वसम्बन्धेन कर्मसम्बन्धेन अस्ति इति दृश्यते। एतत् यथा अनिल महोदयेन दर्शितं तत्र संसाधन्याम् ऑटोमेटिकली भवति। परन्तु कस्य केन सह सम्बन्धः इत्यादिकं मैनुअल इंटरवेंशन अस्ति खलु, तस्य नावीन्यम् अत्र वर्तते। आम् तद् यथा कथञ्चिदपि दातुं शक्यते। भवन्तः अहम् एतत् समभाजयामि, भवन्तः गृहं गत्वा कर्तुं शक्नुवन्ति अवश्यमेव। महोदय तत्र कर्ता कर्म यदस्ति तद् स्वयमेव न आगच्छति, अस्माभिरेव दातव्यम्। अतः यत्किञ्चिदपि दीयते तदागच्छति। वयं यद् दद्मः सत्यम्। इतोपि अन्तिमम् एकं दर्शयित्वा विरमामः, समयः अतीतः एव। अत्र तर्कसङ्ग्रहः इति वयं ग्रन्थं जानीमः एव, प्रसिद्धः ग्रन्थः। अस्य ऑन्टोलॉजिकल रिप्रेजेंटेशन इति कृतमस्ति। ऑन्टोलॉजी नाम सामान्यविशेषभावेन येषां सम्बन्धः, दैट इज कॉल्ड एज ऑन्टोलॉजी। पदार्थः द्रव्यम् इति अस्ति। अतः द्रव्यं नाम किं? द्रव्यं पदार्थः एव। अतः अग्रे गच्छामः। पृथिवी द्रव्यमेव, अतः तत्र सामान्यविशेषभावः सामान्येन द्रव्यम् इति। एवं अत्र लक्षणम् अपि दर्श्यते। द्रव्यम् इति अस्ति, तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि न वैव इति सम्पूर्णं वाक्यं, तर्कसङ्ग्रहवाक्यम् अपि अत्र दर्श्यते। आकाशं शब्दगुणकम् आकाशम् इति सम्पूर्णं लक्षणसहितम् आगच्छति। एवं पाठनार्थम् एतस्य प्रयोजनं भवति इति अस्माकं मतिः। एवमस्ति। अयं प्रक्रमः तु पाठनप्रक्रमः। अत्र किम् अस्ति, कथं तस्य ऑन्टोलॉजिकल रिप्रेजेंटेशन भवति, छात्राणां कृते अस्माभिः कृतम् एतत् एव। अस्तु किन्तु एकवारं पाठयामः तदेव ते तत्र पश्यन्ति चेत् सम्यक् तत् क्लासिफिकेशन् अवगच्छन्ति इति योजयामः। एवम् एवम् एवं कर्तुं शक्यते। प्रिलिमिनरी कृतमस्ति। पुनश्च एतस्य ऑटोमेटिक जनरेशन टूल अपि निर्मितमस्ति। अर्थात् इदानीमेव यदि एवं नूतनं किमपि निर्मातव्यं चेत् अत्रैव लैव् इति गम्यते चेत् साक्षात् XML फॉर्मेट् इति किञ्चित् भवति, तत्र तद् द्वारा दीयते चेत् इदानीमेव नूतनं
एवं निर्मातुं शक्यते. इत्युक्ते इदानीम् एतादृश वेदान्तसारस्य अर्थसङ्ग्रहस्य एतादृशः ग्रन्थाः भवन्ति, तेषामपि एवं कर्तुं शक्यते. तेन छात्राः अवश्यम् अति शीघ्रमेव पठितुं शक्नुवन्ति. इदानीं साफ्ट्वेर् इंजिनियर्स् बहवः आगच्छन्ति अस्माकं सविधे पठनीयमिति. किन्तु एतादृशं ग्रन्थं पाठयामः चेत् बहु कालः भवति, तेषां समयोपि नास्ति, ते किञ्चित् जस्ट् पठितुम् इच्छन्ति. अतः एतादृशम् अस्माभिः एतादृशप्रकल्पाः क्रियन्ते अस्माभिः. नास्ति सत्यं. नास्ति नास्ति अङ्गीकुर्मः एवम् एवम् अङ्गीकुर्मः. सत्यमुक्तम्. अन्यरीत्या कर्तुं शक्यते एतादृश. सत्यं भणितम्. एवम्. इदानीम् अस्माभिः महाभाष्यस्यापि शास्त्र मैपिङ्ग् इति क्रियते. अध्यायत्रयं समाप्तम् एतावता. तदपि इदानीं समयः अभावात् तन्त्रयुक्ति अनुगुणं तस्य विभागादिकं कृत्वा तन्त्रयुक्तिः का भवति इति कृत्वा तदपि एतादृशं क्रियते अस्माभिः महाभाष्ये क्रियते. भवता सत्यं भणितं तत् तथैव भवति. So, thank you. Any questions are there? Mahoday, we have a question here. Yes. It is not a question. I heard Kaviyati. Okay, Yes. fine. Yeah. How Kaviyanaha ityapi shrutam bhavata mukhena bhavataha mukhena. Kadam Kaviyanah? कवियामः. अत्र कवियामः इति अस्ति. कवियामः इति एव, वा न तु कवियानः. नैव नैव समीचीनं नैव. समीचीनं. कवियामः इति. कवियान शत्रु शानजन्तं प्रयुक्तं वा इति नैव. नकारः श्रुतः कवियन. यदि नैव, नैव. भवद्भिः कर्तव्यं चेत् कवियत् इत्येव वक्तव्यं किल. नैव नैव समीचीनं. नैव. समीचीनं. धन्यवादाः. Excellent presentation. धन्यवादाः. Amba madam has. Yes. So I have just small suggestions. This Anvay Chitranam, if you go to Anvay Chitranam, Yes, there some suggestions regarding. Will you please open that one? Yes, I'm just opening. Yeah. Correct. Yeah. Okay. So first thing is the arrows, the way we use arrows and the way you use arrows, there is a difference. See, the arrow head is with anuyogi for us, not with the pratiyogi. Atra kartrutvam nrupe vartate na tu abhute, abhut shabde. Bhu dhatu jo hai, that one denotes the vyapar, and kartrutva is in rupa. Similarly, vibudha sakhaha, parantapaha, all these are the visheshanas of nrupa. So nrupa is not the visheshana. See, when we do the shabda bodha, then in the shabda bodha we have nrupa kartruka. So that bahuvrihi samasa is there. Kartruka we are saying. So nrupa is the karta of such and such activity. Okay, nrupa kartruka bhavana kriya or whatever. Satta. Nrupa kartruka satta you will say. Okay, so we use the arrows in a different direction. That is one observation. Another one, the colors that you are using are different from our colors. Now, why I am pointing out this is, see, there are already different color schemes. Professor Hewitt has one color coding scheme, and we are having another color coding scheme, and you have third different color coding scheme. In the case of heritage splitter, the colors are for the categories. So whether it is a noun or a verb, they have different, he is using different colors. Whereas we are using different colors for different karakas or the relations. And you are also using different colors for different relations. From the student's perspective, I feel that we should have some convergence, some commonality. Otherwise, students will get confused. This is my observation. Of course, we can have discussions on this and we can arrive at
some common colors. This is what we did with Professor Gerard Hewitt's color coding scheme also. So now we are trying to use colors in such a way that they are compatible, so that students don't get much confused. Similarly, here also, I am just suggesting this. Okay, but if student moves from one system to another, he should not find it much difficult. This is the idea. Okay. Thank you very much, ma'am. We actively accept that suggestion. So we will have more discussions and we'll come to a convergence. Sure. Definitely. Sure. But Okay. there is one more point I would like to point out here regarding the arrow direction. So it was a conscious decision that we made. The reason was we wanted the arrow marks to indicate a sentence. For example, Vibudha Sakhaha Nripaha Abhut. Parantapaha Nripaha Abhut. Or for in the second diagram, Swayam Sanatanaha Upagamat. So yeah, this but was our then the relation name. So essentially you have a different convention. Okay. So you may say that in your case, not the arrowhead, but the arrow tail denotes the kartrutva. Okay. Karta is at the arrow tail, not at the arrowhead. Fine, fine. But these will unnecessarily lead to confusion in the mind of a speaker, listener. When one switches from one system to another, they should be then told about that. That's the only. Yeah. Definitely. Fine. Sure. Okay. We'll accept that suggestion. Oh, okay, fine. Thank you. So are all presentations over, or any more presentations are there? Ankit, Hello. Ankit Mishra Hello. is presenting. Listening. You gave yellow color to the word Swayam also. Do you mean it is Karta? It was Kartru Samanadhikaranam. So related to Swayam Sanatana. Mohoday Tatra तत् चर्चनीयः विषयः यतोहि कर्तृसमानाधिकरणम् अस्ति वा न वा इति सः भिन्नः विषयः तदनुगुणम् अस्माभिः वर्णनं कृतम् करेक्ट् वर्णानाम् अभावः महोदय तावन्तः सम्बन्धाः सन्ति अतः वर्णानां तथा नास्ति भवता अयं वर्णः कर्तारं सूचयितुमिति भवतः अभिप्रायः समीचीनम् आम् अनन्तरं कर्तारं सूचयितुम् इत्युक्तौ अन्यानि पदानि दत्तानि स्पष्टतः ज्ञायन्ते इदं पदं कर्तृवाचकमिति but when you had given this color to this word swayam how it is clear you are thinking satyam muktam. So for these words, see, it is not only this word like this so many words would be there for which we have to think again and we have to come to a conclusion. Yes, that is just it's a suggestion for you. Yes, please keep it in our mind and go ahead. We'll do that. Yes. Anyhow, I appreciate your work. Dhanyawad. Excellent. Thank you. Dhanyawada sarvebhyah. Namo namah. There is some suggestion by Prasanna Venkatesh. Yes, Prasanna. Prasanna ji can go ahead. Unmute. Prasanna. Please ask your question. Yes. Okay. So in the interface for the Anvaya, this one, they can instead of giving karta, typing karta, visheshana, etc. If there is a drop-down box, so that it will be easier to map. That is, you give an input, we have the words split, and we have the drop-downs next to it with the predefined relationships, so that it will be easier to select. Even the connection to which word, like 3, 1, 2, etc. Yes. Yeah. Thank you. So we are working on auto completion as well, so that will help. Yes. Okay. Yeah. Thank you. Thank you. Thank you very much. And Ankit is asking one more time he would like to connect. Okay. Do we have time? It's almost 2 o'clock.
Probably he can just show a screenshot of the tool and we can. Yeah. Right. Yeah. So Ankit, please try once again. Ankit, will you please try once again? Ankit, Hoday, can you please do now? You can show a screenshot of your tool. And then later on we can discuss. हेलो, नथिंग इज विजिबल ऑन द स्क्रीन. स्क्रीन पे कुछ भी नहीं दिख रहा है, पूरा ब्लैंक है. Ma'am, I think we can, in the interest of time, we can take this on later via email or so. Sure. Yeah. Thank you, Ankit Mahoday. Ma'am, can we please have some closing remarks from the chair? Yes. So actually, I know that all of you are now hungry. It is almost 2 o'clock. We have already overshoot the time. So the presentations were really very interesting, wide-ranging as well. Right from Kyoko demonstrating the Vedic, the various kinds of relations among various Vedic texts. And then we have other good presentations by both the Karnataka Sanskrit University team as well as Prasanna Venkatesh, a spell checker. Actually, spell checker is very much needed for all of us. And good that young people like Prasanna, who are coming from who are from not from computer science background, but from the Sanskrit background, are coming forward. Same with Ankit. Unfortunately, he was not able to demonstrate the tool, but what he has done is just gives us an idea about or it gives a kind of encouragement to all the master students or the PhD students coming with Sanskrit background, that they can do, they themselves can start writing programs and developing small tools. And once we have these small bricks available, Bhavana Nirmiti is we can expect a good bhavana in a short period of time. So thank you very much for all the very nice presentations by all of you. And I look forward to similar sessions again in the coming World Sanskrit Conference. And also we are planning to have the next International Symposium on Sanskrit Computational Linguistics at Pondicherry in the month of February 2024 we are planning. So I expect all of you to participate in that. And there are many more students who will be interested in participating. So start working towards it, and we look forward to see all of you again in the next demonstration sessions in coming conferences. And thank you very much for giving me opportunity to chair the session. Namaste. Thank you. Thank you very much, ma'am, for the concluding remarks and the guidance provided by you. Thank you. Yeah, we will be closing the session now. So thank you very much.
सर्वेभ्यः आगतेभ्यः विद्वद्भ्यः पुनश्च ये शोधकर्तारः सन्ति यैः अत्र प्रदर्शितं टूल डेमो यैः कृतं सर्वेभ्यः मम प्रणामाः विनिवेद्यन्ते। सर्वेभ्यो नमः। इदानीं भोजनं प्रति वयं गच्छामः। धन्यवादाः। तदनन्तरं सार्धद्विवादने पुनर्मिलामः। अत्र पैरेलल सेशन्स भवन्ति, युगपदेव प्रवर्तन्ते। 2:40 सार्धद्विवादने मास्तु, यतोहि समयस्य अभावः। 3:00 कुर्मः। 2:45 2:45 अस्तु।